இப்போ நாம ஸ்ரீ சிவ மகா புராணம் மூல பாராயணம் பண்ண ஆரம்பிக்க போறோம். அதுல முதலாவது வித்யேஸ்வர சம்ஹிதா. சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயே சர்வ விக்னோபசாந்தயே யஸ்மாத் சர்வம் சமுத்பன்னம் சராசரமிதம் ஜகத் இதம் நமோ நடேசாய தஸ்மை காருண்யமூர்த்தயே குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வர குரு சாட்சாத் பரம் பிரம்ம தஸ்மை ஸ்ரீ குரவே நம ஸ்ரீமத் சிவபுராணாக்ய பிரத்யக்ஷஸ்வம் மகேஸ்வர ஸ்ரவணார்த்தம் ஸ்வீகிருதோதி சந்துஷ்டோ பவ வைமயி மனோரதோ மதீயோயம் கர்த்தவ்ய சஃலஸ்வய நிர்விக்னேன சுகம் பூர்ணம் கதா ஸ்ரவணமஸ்து மே பவாப்திமக்னம் தீனம் மாம் சமுத்தர பவார்ணவாத் கர்ம கிரஹ கிரஹீதாங்கம் தாசோஹம் தவ சங்கர. ஓம். அத பிரதமோத்யாயஹ முனி பிரஸ்னஹ ஆத்யந்த மங்கல மஜாத சமான பாவம் ஆர்யம் தமேஷ மஜராமரமாத்மதேவம் பஞ்சானனம் பிரபல பஞ்ச வினோதசீலம் சம்பாவயே மனசி சங்கரம் அம்பிகேசம். யாச உவாச தர்மக்ஷேத்ரே மஹாக்ஷேத்ரே கங்கா காலிந்தி சங்கமே பிரயாகே பரமே புண்யே பிரம்மலோகஸ்ய வர்த்மணி முனய சம்ஷிதாத்மான ஸ்ருத்ய வ்ரத பராயணாஹ மஹௌஜசோ மஹாபாகா மஹாசத்ரம் விதே நிரே தத்ர சத்ரம் சமாகர்ண்ய வியாச சிஷ்யோ மகாமுனிஹி ஆஜகாம முனீன் த்ரஷ்டும் சூத பௌராணிகோத்தமஹ தம் த்ருஷ்ட்வா சூத மாயாந்தம் ஹர்ஷிதா முனயஸ்ததா சேதசா சுப்ரதன்னேன பூஜாம் சக்ருர்யதா விதி ததோ வினய சம்யுக்தாஹ ப்ரோச்சு சாஞ்சலயச்சதே சுப்ரதன்னா மகாத்மான ஸ்துதிம் க்ருத்வா யதா விதி ரோமஹர்ஷண சர்வஜ்ஞ பவான் வை பாக்ய கௌரவாத் புராண வித்யாமகிலாம் வியாசாத் பிரத்யர்த்தமீவான் தஸ்மாத் ஆச்சரிய பூதானாம் கதானாம் த்வம் ஹி பாஜனம் ரத்னானாம் உருசாரானாம் ரத்னாகார இவார்ணவஹ யச்ச பூதம் ச பவ்யம் ச யச்சான்யத் வஸ்து வர்த்ததே நத்வயா அத்ரிதிதம் கிஞ்சித் த்ரிஷு லோகேஷு வித்யதே த்வம் மதிஷ்டசாதஸ்ய தர்சனார்த்திமிஹாகதஹ குருவன் கிமபி நஸ்ரேயோ நவ்ருதா கந்துமர்ஹசி தத்வம் ஸ்ருதம் ஸ்மனஸ்ஸர்வம் பூர்வமேவ சுபாசுபம் நத்ருப்திம் அதிகச்சாமஹ ஸ்ரவணேச்சா முஹுர்முஹு இதானீமேகமேவாஸ்தி ஸ்ரோதவ்யம் சூதசன்மதே தத்ரஹஸ்யமபி ப்ரூஹி யதி தே அனுக்ரஹோ பவேத் ப்ராப்தே கலியுகே கோரே நராஃ புண்ய விவர்ஜிதாஹ துராச்சாரரதாஃ ஸர்வே சத்யவார்த்தா பராங்முகாஹ பராபவாத நிரதாஹ பரத்ரவ்யாபிலாஷினஹ பரஸ்த்ரீ சக்த மனதஹ பரஹிம்சா பராயணாஹ தேஹாத்ம த்ருஷ்டயோ மூடா நாஸ்திகாஹ பசுபுத்தயஹ மாத்ருபித்ருக்ருதத்வேஷாஹ ஸ்த்ரீதேவாஹ காமகிங்கராஹ விப்ரா லோபக்ரஹ க்ரஸ்தா வேத விக்ரய ஜீவினஹ தனார்ஜனார்த்தம் அப்யஸ்த வித்யா மத விமோஹிதாஹ த்யக்த ஸ்வஜாதி கர்மானஃ ப்ராயஜஹ பரவஞ்சகாஹ த்ரிகால சந்தியாஹீனா ப்ரஹ்ம போத விவர்ஜிதாஹ அதயாஹ பண்டிதம் மன்யாஹ ஸ்வாசார வ்ரதலோபகாஹ கிருஷ்யுத்யமரதா க்ரூரஸ்வபாவா மலினாசயாஹ க்ஷத்ரியாச ததா சர்வே ஸ்வதர்ம த்யாகசீலினஹ அசத்சங்கா பாபரதா வ்யபிசார பராயணாஹ அசூரா அரண பிரீதாஹ பலாயன பராயணாஹ குசௌர வ்ருத்தய சூத்ரஹ காமகிங்கர சேததஹ சஸ்திராஸ்திர வித்யயா ஹீனா தேனு விப்ராவனோந்திதாஹ சரண்யாவனஹீனாஶ்ச காமிஞ்யூதி மிருகாஹ சதா பிரஜா பாலன சத்தர்ம விஹீனா போக தத்பராஹ பிரஜா சம்ஹாரகா துஷ்டா ஜீவஹிம்சாகரா முதா வைஷ்யாஹ சம்ஸ்காரஹீனாதே சுதர்ம த்யாகசீலினஹ குபதாஹ ஸ்வார்ஜனரதா ஸ்தூலா கர்ம குவுர்த்தயஹ குருதேவ த்விஜாதீனாம் பக்திஹீனாஹ குபுத்தயஹ அபோஜித த்விஜாஃ ப்ராய க்ருபணா பத்த முஷ்டயஹ காமினீ ஜார பாவேஷு சுரதா மலினாசயாஹ லோப மோஹ விசேதஸ்காஹ பூர்த்தாதிஷு வ்ருஷோந்திதாஹ தத்வச்சூத்ராஜயே கேசித் ப்ராஹ்மணாச்சார தத்பராஹ உஜ்வலாக்ருதயோ மூடாஹ சுதர்ம த்யாகசீலினஹ கர்த்தாரஸ்தபசாம் பூயோ த்விஜ தேஜோபஹாரகாஹ சிஷ்வல்ப மிருத்யுகாராஶ்ச மந்த்ரோச்சார பராயணாஹ சாலக்ராமசிலாதீனா பூஜகா ஹோம தத்பராஹ
प्रतिकूल विचाराश्च कुटिला द्विजदूषकाः धनवन्धः कुकर्माणो विद्यावन्तो विवादिनः आख्यानोपासना धर्मवक्तारो धर्मलोभकाः सभूपाकृतयो दम्भाः सुदातारो महामदाः विप्रादीन् सेवकान् मत्वा मन्यमाना निजम् प्रभुम् स्वधर्मरहिता मूढाः शङ्कराः क्रूरबुद्धयः महाभिमानिनो नित्यम् चतुर्वर्णविलोपकाः सुकुलीनान्निजान्मत्वा चतुर्वर्णैर्विवर्तनाः सर्ववर्णभ्रष्टकरा मूढाः सत्कर्मकारिणः श्रियश्च प्रायशो भ्रष्टा भर्तृवज्ञानकारिकाः स्वशुरद्रोहकारिण्यो निर्भया मलिनासनाः कुहावभावनिरताः कुशीला स्मरविह्वलाः जारसङ्गरता नित्यम् स्वस्वामि विमुखास्तथा तनया मातृपित्रोश्च भक्तिहीना दुराचयाः अविद्यापाठका नित्यम् रोगग्रसितदेहकाः एतेषाम् नष्टबुद्धीनाम् स्वधर्मत्यागशीलिनाम् परलोकेऽपि हलोके कथम् सूतगतिर्भवेत् इति चिन्ताकुलम् चित्तम् जायते सततम् हिनः परोपकारसदृशो नास्ति धर्मोऽपरः खलु लघूपायेन येनैषाम् भवेत् सद्योघनाशनम् सर्वसिद्धान्ततद्वित्वम् हि कृपया तद्वदाधुना व्यास उवाच इत्याकर्ण्यवचस्तेषा मुनीनाम् भावितात्मनाम् मनसा शङ्करम् स्मृत्वा सूतः प्रोवाच तान्मुनीन् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् मुनिप्रश्नवर्णनम् नाम प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः ओम्। ओम् मुनिप्रश्नानुरुत्तराणि सूत उवाच साधुपृष्टम् साधवो वस्त्रैलोक्यहितकारकम् गुरुम् स्मृत्वा भवत्स्नेहाद्वक्ष्येतच्छृणुतादरात् वेदान्तसार सर्वस्वम् पुराणम् चैवमुत्तमम् सर्वाघौघोद्धरकरम् परत्र परमार्थदम् कलिकल्मष विध्वंसि यस्मिन् शिवयशः परम् विजृम्भते सदा विप्राम् चतुर्वर्गफलप्रदम् तस्याध्ययनमात्रेण पुराणस्य द्विजोत्तमाः सर्वोत्तमस्य शैवस्य ते यास्यन्ति सुसद्गतिम् तावद्विजृम्भते पापम् ब्रह्महत्या पुरःसरम् यावच्छिवपुराणम् हि नोदेष्यति जगत्यहो तावत्कलिमहोत्पाताः सञ्चरिष्यन्ति निर्भयाः यावच्छिवपुराणम् हि नोदेष्यति जगत्यहो तावत्सर्वाणि शास्त्राणि विवदन्ते परस्परम् यावच्छिवपुराणम् हि नोदेष्यति जगत्यहो तावत्स्वरूपम् दुर्बोधम् शिवस्य महतामपि यावच्छिवपुराणम् हि नोदेष्यति जगत्योः तावद्यमभटाक्रूराः सञ्चरिष्यन्ति निर्भयाः यावच्छिवपुराणम् हि नोदेष्यति जगत्योः तावत्सर्वपुराणानि प्रगर्जन्ति महीतले यावच्छिवपुराणम् हि नोदेष्यति जगत्योः तावत्सर्वाणि तीर्थानि विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति जगत्योः तावत्सर्वे मुदा मन्त्रा विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले तावत्सर्वाणि क्षेत्राणि विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले तावत्सर्वाणि पीठानि विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले तावत्सर्वाणि दानानि विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले तावत्सर्वे च ते देवा विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले तावत्सर्वे च सिद्धान्ता विवदन्ते महीतले यावच्छिवपुराणम् हि नोदेष्यति महीतले अस्य शैवपुराणस्य कीर्तनश्रवणाद्विजाः फलम् वक्तुम् न शक्नोमि कार्त्स्न्येन मुनिसत्तमाः तथापि तस्य माहात्यम् वक्ष्ये किञ्चित् तु ओ नघाः चित्तमाधाय शृणुत व्यासेनोक्तम् पुरा मम एतच्छिवपुराणम् हि श्लोकम् श्लोकार्धमेव च यः पठेद्भक्तिसंयुक्तः स पापान्मुच्यते क्षणात् एतच्छिवपुराणम् हि यः प्रत्यहमदन्द्रितः यथाशक्ति पठेद्भक्त्यात् स जीवन्मुक्त उच्यते एतच्छिवपुराणम् हि यो भक्त्यार्चयते सदा दिने दिने अश्वमेधस्य फलम् प्राप्नोत्यसंशयम् एतच्छिवपुराणम् यः साधारणपदेच्छया अन्यत शृणुयात् सोऽपि मत्तो मुच्येत पादकात् एतच्छिवपुराणम् यो नमस्कुर्यात् अदूरतः सर्वदेवार्चनफलम् स प्राप्नोति न संशयः एतच्छिवपुराणम् वै लिखित्वा पुस्तकम् स्वयम् यो दद्या शिवभक्तेभ्यस्तस्य पुण्यफलम् शृणु
अधीतेषु च शास्त्रेषु वेदेषु व्याकृतेषु च यत्फलम् दुर्लभम् लोके तत्फलम् तस्य सम्भवेत् एतत् शिवपुराणम् हि चतुर्दश्याम् उपोषितः शिवभक्तसभायाम् यो व्याकरोति स उत्तमः प्रत्यक्षरम् तु गायत्री पुरश्चर्या फलम् लभेत् ह्यभुक्त्वा किलान् कामानन्दे निर्वाणताम् व्रजेत् उपोषितश्च दुर्दश्याम् रात्रौ जागरणान्वितः यः पठे शृणुयाद्वापि तस्य पुण्यम् वदाम्यहम् कुरुक्षेत्रादि निखिल पुण्यतीर्थेष्वनेकजः आत्मतुल्यधनम् सूर्यग्रहणे सर्वतो मुखे विप्रेभ्यो व्यासमुखेभ्यो दत्त्वा यत्फलमश्नुते तत्फलम् सम्भवेत्तस्य सत्यम् सत्यम् न संशयः एतच्छिवपुराणम् हि गायते योऽप्यहर्निधम् आज्ञाम् तस्य प्रतीक्षेरन् देवा इन्द्रपुरोगमाः एतच्छिवपुराणम् यः पठन् शृण्वन् हि नित्यजः यद्यत् करोति सत्कर्म तत्कोटिगुणितम् भवेत् समाहितः पठेद्यस्तु तत्र श्रीरुद्रसंहिताम् स ब्रह्मग्नोऽपि पूतात्मा त्रिभिरेव दिनैर्भवेत् ताम् रुद्रसंहिताम् यस्तु भैरव प्रतिमान्दिके त्रिः पठेत् प्रत्यहम् मौनी सकामानखिलान् लभेत् ताम् रुद्रसंहिताम् यस्तु सम्पठेत् वटबिल्वयोः प्रदक्षिणाम् प्रकुर्वाणो ब्रह्महत्या निवर्तते कैलाससंहिता तत्र ततोऽपि परमास्मृता ब्रह्मस्वरूपिणी साक्षा प्रणवार्थप्रकाशिका कैलाससंहितायास्तु माहात्म्यम् वेत्ति शङ्करः कृष्णम् तदर्थम् व्यासश्च तदर्थम् वेद्यहम् द्विजाः तत्र किञ्चित् प्रवक्ष्यामि कृष्णम् वक्तुम् न शक्यते यज्ञात्वा तत्क्षणाल्लोकश्चित्तशुद्धिमवाप्नुयात् न नाशयति तद्यत्पापम् सारौद्रीसंहिता द्विजाः तन्न पश्याम्यहम् लोके मार्गमानोऽपि सर्वदा शिवेनोपनिषत्सिन्धुमन्थनोत्पादिता मुदा कुमारायार्पिताम् ताम् वै सुधाम् पीत्वा मरो भवेत् ब्रह्महत्यादिपापानाम् निष्कृतिम् कर्तुमुद्यतः मासमात्रम् संहिताम् ताम् पठित्वा मुच्यते ततः दुष्प्रतिग्रह दुर्भोज्य दुरालापादिसम्भवम् पापम् सकृत्कीर्तनेन संहिता सा विनाशयेत् शिवालये बिल्भवने संहिताम् ताम् पठेत्तु यः स यत्फलमवाप्नोति तद्वाचोऽपि न गोचरे संहिताम् ताम् पठन् भक्त्या यः श्राद्धे भोजये द्विजान् तस्य ये पितरः सर्वे यान्ति शम्भोः परम् पदम् चतुर्दश्या निराहारो यः पठेत् संहिताम् च ताम् बिल्वमूले शिवः साक्षात् सदेवैश्च प्रपूज्यते अप्यन्याः संहितास्तत्र सर्वकामफलप्रदाः उभे विशिष्टे विज्ञेये लीला विज्ञानपूरिते तदिदम् शैवमाख्यातम् पुराणम् वेदसंहितम् निर्मितम् तच्छिवेनैव प्रथमम् ब्रह्मसंहितम् विद्येशम् च तथा रौद्रम् वैनायकम् अथौमिकम् मात्रम् रुद्रैकादशकम् कैलासम् शतरुद्रकम् कोटिरुद्रसहस्राद्यम् कोटिरुद्रम् तथैव च वायवीयम् धर्मसंज्ञम् पुराणम् इति भेददः संहिता द्वादशमिता महापुण्यतरा मताः तासाम् सङ्ख्याम् ब्रुवे विप्राः शृणुतादरतोऽखिलम् विद्येशम् दशसाहस्रम् रुद्रम् वैनायकम् तथा औमम् मातृपुराणाज्ञम् प्रत्येकाष्टसहस्रकम् त्रयोदशसहस्रम् हि रुद्रैकादशकम् द्विजाः षट्सहस्रम् तु कैलासम् शतरुद्रम् तदर्थकम् कोटिरुद्रम् त्रिगुणितम् एकादशसहस्रकम् सहस्रकोटिरुद्राख्यम् उदितम् ग्रन्थसङ्ख्यया वायवीयम् खाब्दिशतम् धर्मम् रविसहस्रकम् तदेवम् लक्षसङ्ख्याकम् शैवसङ्ख्याविभेदतः व्यासेन तत्तु संक्षिप्तम् चतुर्विंशत्सहस्रकम् शैवम् तत्र चतुर्थम् वै पुराणम् सप्तसंहितम् शिवे सङ्कल्पितम् पूर्वम् पुराणम् ग्रन्थसङ्ख्यया शतकोटिप्रमाणम् हि पुरा सृष्टौ सुविस्तृतम् यस्तेष्टादशभाजैव पुराणे द्वापरादिषु चतुर्लक्षेण संक्षिप्ते कृते द्वैपायनादिभिः प्रोक्तम् शिवपुराणम् हि चतुर्विंशत्सहस्रकम् श्लोकानाम् सङ्ख्यया सप्तसंहितम् ब्रह्मसंहितम् विद्येश्वराख्या तत्राद्या रौद्री ज्ञेया द्वितीयिका तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका पञ्चमी चैव सौम्याख्या षष्ठी कैलाससंज्ञिका सप्तमी वायवीयाख्या सप्तैवम् संहिता मताः ससप्तसंहितम् दिव्यम् पुराणम् शिवसंज्ञकम् वरीवर्ति ब्रह्मतुल्यम् सर्वोपरिगतिप्रदम् एतच्छिवपुराणम् हि सप्तसंहितमादरात् परिपूर्णम् पठेद्यस्तु स जीवन्मुक्त उच्यते हृतिस्मृतिपुराणेतिहासागमशतानि च एतच्छिवपुराणस्य नार्हन्त्यल्पाम् कलामपि
शैवं पुराणममलं शिवकीर्तितं तत् व्यासेन शैव प्रवनेन च संगृहीतं संक्षेपतः सकल जीव गुणोपकारं तापत्र यज्ञमतुलं शिवदं सतां हि निकैतवो धर्म इह प्रगीतो वेदांत विज्ञानमयः प्रधानः अमत्सरान्तर्बुधवेद्यवस्तु सत्संक्लुप्तं मन्त्रौघत्रिवर्गयुक्तं शैवं पुराणतिलकं खलु सत्पुराणं वेदान्तवेद विलसत् परवस्तु गीतं यो वै पठे च शृणुयात् परमादरेण शम्भुप्रियः स हि लभेत् परमां गतिं वै इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां तृतीयः ओम् तत्सत्। अथ तृतीयोऽध्यायः साध्यसाधनविचारः। ओम् व्यास उवाच इत्याकर्ण्यवचः सौतम् प्रौचुस्ते परमर्षयः वेदान्तसार सर्वस्वम् पुराणम् श्रावयाद्भुतम् इति श्रुत्वा मुनीनाम् स वचनम् सुप्रहर्षितः संस्मरन् शङ्करम् सूतः प्रोवाच मुनिसत्तमान् सूत उवाच शृण्वन्दुर्षयः सर्वे स्मृत्वा शिवमनामयम् पुराणप्रवनम् शैवम् पुराणम् वेदसारजम् यत्र गीतम् त्रिकम् प्रीत्या भक्तिज्ञानविरागकम् वेदान्तवेद्यम् तद्वस्तु विशेषेण प्रवर्णितम् सूत उवाच शृण्वन्दुर्षयः सर्वे पुराणम् वेदसारजम् पुराकालेन महता कल्पेऽतीते पुनः पुनः अस्मिन्नुपस्थिते कल्पे प्रवृत्ते सृष्टिकर्मणि मुनीनाम् षट्कुलीनानाम् ब्रुवतामितरेतरम् इदम् परमिदम् नेति विवादः सुमहानभूत् तेऽभिजग्मुर्विधातारम् ब्रह्मानम् प्रष्टुमव्ययम् वाग्भिर्विनय गर्भाभिः सर्वैः प्राञ्जलयो ब्रवन् त्वम् हि सर्वजगद्धाता सर्वकारणकारणम् कः पुमान् सर्वतत्त्वेभ्यः पुराणः परतः परः ब्रह्मोवाच यतो वाचो निवर्तन्ते अप्राप्य मनसा सह यस्मात् सर्वमिदम् ब्रह्म विष्णुरुद्रेन्द्रपूर्वकम् साहूतेन्द्रियै सर्वैः प्रथमम् सम्प्रसूयते एष देवो महादेवः सर्वज्ञो जगदीश्वरः अयम् तु परया भक्त्या दृश्यते नान्यथा क्वचित् रुद्रो हरिर्हरश्चैव तथान्ये च सुरेश्वराः भक्त्या परमया तस्य नित्यम् दर्शनकाङ्क्षिणः बहुनात्र किमुक्तेन शिवे भक्त्या विमुच्यते प्रसादा देवता भक्तिः प्रसादो भक्तिसम्भवः यतेहाङ्कुरतो बीजम् बीजतो वा यथाङ्कुरः तस्मादीश प्रसादार्थम् यूयम् गत्वा भुवम् द्विजाः दीर्घदत्रम् समाकृध्वम् यूयम् वर्षसहस्रकम् अमुष्यैवाध्वरेशस्य शिवस्यैव प्रसादतः वेदोक्तविद्यासारम् तु जायते साध्यसाधनम् मुनय ऊचुः अथ किम् परमम् साध्यम् किम् वा तत्साधनम् परम् साधकः कीदृशस्तत्र तदिदम् ब्रूहि तत्त्वतः ब्रह्मोवाच साध्यम् शिवपदप्राप्तिसाधनम् तस्य सेवनम् साधकस्तत्प्रसादाद्यो नित्यादिफलनिःस्पृहः कर्म कृत्वा तु वेदोक्तम् तदर्पितमहाफलम् परमे च पदप्राप्तिः सालोक्यादिकम् क्रमाततः तत्तद्भक्त्यनुसारेण सर्वेषाम् परमम् फलम् तत्साधनम् बहुविधम् साक्षादीशेन बोधितम् संक्षिप्य तत्र वत्सारम् साधनम् प्रब्रवीम्यहम् श्रोत्रेण श्रवणम् तस्य वचसा कीर्तनम् तथा मनसा मननम् तस्य महासाधनमुच्यते श्रोतव्यः कीर्तितव्यश्च मन्तव्यश्च महेश्वरः इति श्रुतिः प्रमाणम् नः साधनेनामुना परम् साध्यम् व्रज सर्वार्थसाधनैकपरायणः प्रत्यक्षम् चक्षुषा दृष्ट्वा तत्र लोकः प्रवर्तते अप्रत्यक्षम् हि सर्वत्र ज्ञात्वा श्रोत्रेण चेष्टते तस्मात् श्रवणमेवादौ श्रुत्वा गुरुमुखाद्भुतः ततः संसाधयेत् अन्यत् कीर्तनम् मननम् सुधीः क्रमान् मरणपर्यन्ते साधनेऽस्मिन् सुसाधिते शिवयोगो भवेत्तेन सालोक्यादिक्रमाचनैः सर्वाङ्गव्याधयः पश्चात् सर्वानन्दश्च लीयते अभ्यासात् क्लेशमेतद्वै पश्चात् आद्यन्तमङ्गलम् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् साध्यसाधनखण्डे तृतीयोऽध्यायः। ओम्। अथ चतुर्थोऽध्यायः श्रवणकीर्तनमननानाम् श्रेष्ठत्वम्। मुनय ऊचुः मननम् कीदृशम् ब्रह्मन् श्रवणम् चापि कीदृशम् कीर्तनम् वा कथम् तस्य कीर्तयैदद्यथा यथम्। ब्रह्मोवाच पूजा जपेश गुणरूपविलासनाम्नाम् युक्तिप्रियेण मनसा परिशोधनम् यत् तत्सन्ततम् मननमीश्वरदृष्टिलभ्यम् स
सर्वेषु साधनवरेषु विमुख्यमुख्यम् गीतात्मना श्रुतिपदेन च भाषया वा शम्भुप्रतापगुणरूपविलासनाम्नाम् वाचा स्फुटम् तु रसवत्स्तवनम् यदस्य तत्कीर्तनम् भवति साधनमत्र मध्यम् येनापि केन करणेन च शब्दपुञ्जम् यत्र क्वचित् शिवपरम् श्रवणेन्द्रियेण श्रीकेलिव दृढतरम् प्रणिधीयते यत्तद्वै बुधाः श्रवणमत्र जगत्प्रसिद्धम् सत्सङ्गमेन भवति श्रवणम् पुरस्तात् सङ्कीर्तनम् पशुपतेरतदृढम् स्यात् सर्वोत्तमम् भवति तन्मननम् ददन्ते सर्वम् हि सम्भवति शङ्करदृष्टिपाते सूत उवाच अस्मिन् साधनमाहात्म्ये पुरावृत्तम् मुनीश्वराः युष्पदर्थम् प्रवक्ष्यामि शृणुध्वम् अवधानतः पुरा मम गुरुर्व्यासः पराशरमुने श्रुतः तपश्चचार सम्भ्रान्तः सरस्वत्यास्तटे शुभे गच्छन्यदृच्छया तत्र विमानेनार्करोचिषा सनत्कुमारो भगवान् तदर्श मम देशिकम् ध्यानारूढ प्रबुद्धोऽसौ तदर्श तमजात्मजम् प्रणिपत्याः सम्भ्रान्तः परम् कौतूहलम् मुनिः तत्त्वार्घ्यम् अस्मै प्रददौ देवयोग्यम् च विष्टरम् प्रसन्नः प्राहतम् प्रत्वम् प्रभुर्गम्भीरया गिरा सनत्कुमार उवाच सत्यम् वस्तु मुने दद्भ्याः साक्षात्करणगोचरः स शिवोऽथा सहायोऽत्र तपश्चरसि किम् कृते एवमुक्तः कुमारेण प्रोवाच स्वाशयम् मुनिः धर्मार्थकाममोक्षाश्च वेदमार्गे कृतादराः बहुधा स्थापिता लोके मया त्वत्कृपया तथा एवम् भूतस्य मेऽप्येवम् गुरुभूतस्य सर्वदः मुक्तिसाधरकम् ज्ञानम् नोदेति परमाद्भुतम् तपश्चरामि मुक्त्यर्थम् न जाने तत्र कारणम् इत्थम् कुमारो भगवान् व्यासेन मुनिना स्थितः समर्थः प्राह विप्रेन्द्रा निश्चयम् मुक्तिकारणम् श्रवणम् कीर्तनम् शम्भोर्मननम् च महत्तरम् त्रयम् साधनमुक्तम् च विद्यते वेदसम्मतम् पुराहम् अधसम्भ्रान्तो यन्यसाधनसम्भ्रमः अचले मन्दरे शैले तपश्चरणमाचरम् शिवाज्ञया ततः प्राप्तो भगवान्नन्दिकेश्वरः तमे दयालुर्भगवान् सर्वसाक्षी गणेश्वरः उवाच मह्यम् सस्नेहम् मुक्तिसाधनमुत्तमम् श्रवणम् कीर्तनम् शम्भोर्मननम् वेदसम्मतम् त्रिकम् च साधनम् मुक्तो शिवेन मम भाषितम् श्रवणादित्रिकम् ब्रह्मन् कुरुष्वेति मुहुर्मुहुः एवमुक्त्वा ततो व्यासम् सानुगो विधिनन्दनः जगाम स्वविमानेन पदम् परमशोभनम् एवम् मुक्तम् समासेन पूर्ववृत्तान्तमुत्तमम् ऋषयवूचुः श्रवणादित्रयम् सूत मुक्त्युपायस्त्वयेरितः श्रवणादित्रिके शक्तः किम् कृत्वा मुच्यते जनः अयत्नेनैव मुक्तिः स्यात् कर्मणा केन हेतुना इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् साध्यसाधनखण्डे चतुर्थोऽध्यायः ॐ अथ पञ्चमोऽध्यायः शिवलिङ्गमहिमा सूत उवाच श्रवणादित्रिके अशक्तो लिङ्गम् वेरम् च शाङ्करम् संस्थाप्य नित्यमभ्यर्च्य तरेत् संसारसागरम् अपि द्रव्यम् वहेदेव यथा बलम् अवञ्चयन् अर्पयेल्लिङ्गवेरार्थम् अर्चयेद् अपि तन्ततम् मण्डपम् गोपुरम् तीर्थम् मठम् क्षेत्रम् तथोत्सवम् वस्त्रम् गन्धम् च माल्यम् च धूपम् दीपम् च भक्तितः विविधान्नम् च नैवेद्यम् अपूपव्यञ्जनैर्युतम् छत्रम् ध्वजम् च व्यजनम् चामरम् चापि साङ्गकम् राजोपचारवत्सर्वम् धारये लिङ्गवेरयोः प्रदक्षिणाम् नमस्कारम् यथा शक्तिजपम् तथा आवाहनादिसर्गान्तम् नित्यम् कुर्यासु भक्तितः इत्थम् अभ्यर्चयन् देवम् लिङ्गे देरे च शाङ्करे सिद्धिमेति शिवप्रीत्या हित्वापि श्रवणादिकम् लिङ्गवेरार्चनामात्रान्मुक्ताः पूर्वे महाजनाः मुनय ऊचुः देरमात्रे तु सर्वत्र पूज्यन्ते देवतागणाः लिङ्गे देरे च सर्वत्र कथम् सम्पूज्यते शिवः सूत उवाच अहो मुनीश्वराः पुण्यम् प्रश्नमेतन्महाद्भुतम् अत्र वक्ता महादेवो नान्योऽस्ति पुरुष क्वचित् शिवेनोक्तम् प्रवक्ष्यामि कर्मात् गुरुमुखाश्रितम् शिवैको ब्रह्मरूपत्वा निष्कलः परिकीर्तितः रूपित्वात् सकलस्तद्वत् तस्मात् सकलनिष्कलः निष्कलत्वा निराकारम् लिङ्गम् तस्य समागतम् सकलत्वा तथा भेरम् साकारम् तस्य सङ्गतम् सकलाकलरूपद्वात् ब्रह्मशब्दाभिधः परः अपि लिङ्गे च भेरे च नित्यमभ्यर्जते जनैः
अब्रह्मत्वादन्येषां निष्कलत्वं न हि क्वचित् तस्माते निष्कले लिंगे नाराध्यन्ते सुरेश्वराः अब्रह्मत्वाद जीवत्वादधान्ये देवता गणाः तूष्णीं सकलमात्रत्वादर्च्यते वेरमात्रके जीवत्वं शंकराण्येषा ब्रह्मत्वं शंकरस्य च वेदान्तसार संसिद्धं प्रवणा प्रणवार्ते प्रकाशनम् एवमेव पुरा पृष्टो मन्दरे नन्दिकेश्वरः सनत्कुमार मुनिना ब्रह्मपुत्रेण धीमता सनत्कुमार उवाच शिवान्यदेव वंश्यानां सर्वेषाम् अपि सर्वदः वेरमात्रं च पूजार्थं श्रुतं दृष्टं च भूरिजः शिवमात्रस्य पूजायां लिंगं वेरं च दृश्यते अतस्तद्ब्रूहि कल्याणतत्त्वं मे साधुबोधनं नन्दिकेश्वर उवाच अनुत्तरमिमं प्रश्नं रहस्यं ब्रह्मलक्षणं कथयामि शिवेनोक्तं भक्तियुक्तस्य तेन घ शिवस्य ब्रह्मरूपत्वा निष्कलत्वाच निष्कलं लिंगं तस्यैव पूजायां सर्ववेदेषु सम्मतं तस्यैव सकलत्वाच तथा सकलनिष्कलं सकलं च तथा वेरं पूजायां लोकसम्मतं शिवान्येषां च जीवत्वात् सकलत्वाच सर्वतः वेरमात्रं च पूजायां सम्मतं वेदनिर्णये स्वाभिर्भावे च देवानां सकलं रूपमेव हि शिवस्य लिंगं वेरं च दर्शने दृश्यते खलु सनत्कुमार उवाच उक्तं त्वया महाभागलिङ्गभेरप्रचारणं शिवस्य च तदन्येषां विभज्य परमार्थतः तस्मादेव परमं लिङ्गभेरादिसम्भवं श्रोतुमिच्छामि योगीन्द्र लिङ्गाविर्भावलक्षणं नन्दिकेश्वर उवाच शृणुवत्स भवत्प्रीत्या वक्ष्यामि परमार्थतः पुराकल्पे महाकाले प्रपन्ने लोकविश्रुते अयुध्यता महात्मानो ब्रह्मविष्णु परस्परम् तयोर्मानं निराकर्तुं तन्मध्ये परमेश्वरः निष्कलस्तम्भरूपेण स्वरूपं समदर्शयत् तदस्वलिङ्गचिह्नत्वात् स्तम्भनो स्तम्भतो निष्कलं शिवः स्वलिङ्गं दर्शयामास जगतां हितकाम्ययां तदा प्रभृति लोकेषु निष्कलं लिङ्गमैश्वरं सकलं च तथा वेरं शिवस्यैव प्रकल्पितम् शिवान्येषां तु देवानां वेरमात्रं प्रकल्पितं तत्तद्वेरं तु देवानां तत्तद्भोगप्रदं शुभं शिवस्य लिङ्गभेरत्वं भोगमोक्षप्रदं शुभम् इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां पञ्चमोऽध्यायः ॐ अथ षष्ठोऽध्यायः परस्परम् ईश्वरत्वाभिमानिनो विष्णुब्रह्मणोर्युद्धे क्षिप्तपाशुपतास्त्रभीतानाम् अमरानां कैलासयात्रा नन्दिकेश्वर उवाच पुरा कदाचिद् योगीन्द्र विष्णुर्विषधरासनः सुष्वापपरया भूत्या स्वानुगैरपि संमृदः यदृच्छयागतस्तत्र ब्रह्मा ब्रह्मविदाम्बरः अपृच्छत् पुण्डरीकाक्षं शयानं सर्वसुन्दरं तस्त्वं पुरुषवच्छेषे दृष्ट्वा मामपि तृप्तवत् उत्तिष्ठवत्स मां पश्य तव नाथमिहागतम् आगतं गुरुमाराध्यं दृष्ट्वा यो दृप्तवच्चरेत् द्रोहिणस्तस्य मूढस्य प्रायश्चित्तं विधीयते इति श्रुत्वा वचः क्रुद्धो बहिः शान्तवदाचरन् स्वस्ति ते स्वागतं वत्स तिष्ठपीठमिदो विष किमु ते व्यग्रद्वक्त्रं विभाति विषमेक्षणं ब्रह्मोवाच वत्स विष्णो महामानमागतं कालवेगतः पितामहश्च जगद पाता च तव वत्सक विष्णुरुवाच मत्स्थं जगदिदं वत्स मनुषे त्वं हि चोरवत् मन्नाभिकमला जातः पुत्रस्त्वं भाषसे वृथा नन्दिकेश्वर उवाच एवं हि विवदतोस्तत्र मुग्धयोरजयोस्तदा अहमेव वरो न त्वम् अहं प्रभुरहं प्रभुः परस्परं हन्तुकामौ जक्रतुः समरोद्यमं ययुधातेमरौ वीरौ हंसपक्षीन्द्रवाहनौ वैरञ्च्या वैष्णवाश्चैवं यथो युधिरे तदा तावद्विमानगतयः सर्वा वै देवजातयः दिदृक्षवः समाजग्मुः समरं तं महाद्भुतं क्षिपन्तः पुष्पवर्षाणि पश्यन्तः स्वैरमम्बरे सुपर्णवाहनस्तत्र क्रुद्धो वै ब्रह्मवक्षसि उमोच बाणानसहान् अस्त्रां च विविधान् बहून् उमोचाधविधि क्रुद्धो विष्णोरसिदुःसहान् बाणान् अनलसङ्काशानस्त्रां च बहुशस्तदा तदाश्चर्यमिति स्पष्टं तयोः समरगोचरं समीक्ष्य दैवदगणाः दशंशुर्भृशमाकुलाः ततो विष्णु ससंक्रुद्धः श्वसन्त्यसनकर्षितः माहेश्वरास्त्रं मतिमान् सन्दधे ब्रह्मणोपरि ततो ब्रह्मा भृशं क्रुद्धः कम्पयन् विश्वमेव हि
अस्त्रं पाशुपदं घोरं संदधे विष्णुवक्षसि ततस्तदुत्थितं व्योम्नि तपनायुधसन्निभं सहस्रमुखमत्युग्रं चण्डवादभयङ्करं अस्त्रद्वयमिदं तत्र ब्रह्मविष्णोर्भयङ्करम् इत्थं बभूव सुमरं ब्रह्मविष्णोः परस्परं ततो देवगणाः सर्वे विषण्णा भृजमाकुलाः ऊचुः परस्परं तात राजक्षोभे यथा द्विजाः सृष्टिस्थितिश्च संहारस्थिरोभावोऽप्यनुग्रहः यस्मात्र वर्तते तस्मै ब्रह्मणे च त्रिशूलिने अशक्यम् अन्यैर्पदनुग्रहम् विना तृणक्षयोऽप्यत्र यदृच्छया क्वचित् इति देवाभयम् कृत्वा विचिन्वन्तः शिवक्षयम् जग्मुः कैलासशिखरम् यत्रास्ते चन्द्रशेखरः दृष्ट्वैवम् अमराहृष्टाः पदम् तत्पारमेश्वरम् प्रणेमुः प्रणवाकारम् प्रविष्टास्तत्र सद्मनि तेऽपि तत्र सभामध्ये मण्डपे मणिविष्टरे विराजमानमुमया ददृशुर्देवपुङ्गवम् सव्योत्तरेतरपदम् तदर्पितकराम्बुजम् स्वगणैः सर्वतो जुष्टम् सर्वलक्षणलक्षितम् वीज्यमानम् विशेषज्ञैः स्त्रीजनैस्तीव्रभावनैः शंस्यमानम् सदा वेदैरनुगृह्णन्तमीश्वरम् दृष्ट्वैवम् ईशममराः सन्तोषसलिले क्षणाः दण्डवद्दूरतो वत्स नमश्चक्रुर्महागणाः तानवेक्ष्यपदिर्देवान् समीपे चाह्नयद्गणैः अथ संह्लादयन् देवान् देवो देवशिखामणिः अवोचद् अधगम्भीरम् वचनम् मधुमङ्गलम् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् षष्ठोऽध्यायः ओम् अथ सप्तमोऽध्यायः समरे शम्भोरनलस्तम्भाविर्कारः ईश्वर उवाच वत्सका स्वस्ति वः कश्चित् वर्तते मम शासनात् जगच्च देवता वंशः स्वस्वकर्मणि किम् न वा प्रागेव विदितम् युद्धम् ब्रह्म विष्णोर्मया सुराः भवताम् अभितापेन पौनरुक्तेन भाषितम् इति सत्स्मितया माध्व्या कुमार परिभाषया समतोषयदम्बायाः सपदिस्तत्सुरव्रजम् अथ युद्धाङ्गनम् गन्तुम् हरिधात्रोरधीश्वरः आज्ञापयद्गणेशानाम् शतम् तत्रैव संसदि ततो वाद्यम् बहुविधम् प्रयानाय परेचितुः गणेश्वराय सन्नद्धा नानावाहनभूषणाः प्रणवाकारमाद्यन्तम् पञ्चमण्डलमण्डितम् आरुरोहरथम् भद्रम् अम्बिकापतिरीश्वरः ससूनुगणमिन्द्राद्याः सर्वे अनुययुः सुराः चित्रध्वज यजनचामरपुष्पवर्ष सङ्गीतनृत्य निवहैरपि वाद्यवर्गैः सम्मानितः पशुपतिः परया च देव्या साकम् तयोः समरभूमिम् मगात्स सैन्यः समीक्षतु तयोर्युद्धम् निगूढोऽभ्रम् समासितः समाप्तवाद्य निर्घोषः शान्तोरुगणनिःस्वरः अथ ब्रह्माच्युतौ वीरौ हन्तुकामौ परस्परम् माहेश्वरेण शास्त्रेण तथा पाशुपतेन च अस्त्रज्वालिरथो दग्धम् ब्रह्मविष्णोर्जगत्त्रयम् ईशोपितम् निरीक्ष्याथ चकालप्रलयम् भृशम् महानलस्तम्भ विभीषणाकृतिर्बभूव तन्मध्यतले स निष्कलः ते अस्त्रे चापि सज्ज्वाले लोकसंहरणक्षमे निपेतदुक्षणेनैव याविर्भ्यूते महानलेम् दृष्ट्वा तदद्भुतम् चित्रम् अस्त्रशान्तिकरम् शुभम् किमेतद् अद्भुताकारम् इत्यूचुश्च परस्परम् अतीन्द्रियमिदम् स्तम्भम् अग्निरूपम् किमुत्थितम् अस्योर्ध्वम् अपि चाधश्च आवयोर्लक्ष्यमेव हि इति व्यवस्थितौ वीरौ मीलितौ वीरमानिनौ तत्परौ तत्परीक्षा सम्प्रतस्थातेऽथ तत्परम् आवयोर्मिश्रयोश्चत्र कार्यमेकम् न सम्भवेत् इत्युक्त्वा शूकरतनुर्विष्णुस्तस्यादिभीमान् तथा ब्रह्माहंसतनुस्तदन्तम् वीक्षितुम् ययौ भित्त्वा पातालनिलयम् गत्वा दूरतरम् हरिः नापश्यत्तस्य संस्थानम् स्तम्भस्थानलवर्चतः श्रान्तः शूकरहरिः प्राप पूर्वम् रणाङ्गनम् अदगच्छंस व्योम्ना च विधिस्तातपिता तव तदर्श केतके पुष्पम् किञ्चिद्विच्युतमद्भुतम् अतिसौरभ्यमम्लानम् बहुवर्षच्युतम् तथा अन्वीक्ष्य च तयो कृत्यम् भगवान् परमेश्वरः परिहासम् तु कृतवान् कम्पनाचलितम् शिरः तस्मातावनुगृह्णातुम् च्युतम् केतकमुत्तमम् किम् त्वम् वदसि पुष्पेश पुष्पराट्केन वेधृतः आदिमस्याप्रमेयस्त्वम् स्तम्भमभ्याच्युतिश्चिरम् न सम्पश्यामि तस्मात् त्वम् जह्याशाम् अन्तदर्शने अस्यान्तस्य च सेवार्थम् हंसमूर्तिरिवाहिहागतः इतः परम् सखेमेद्य त्वया कर्तव्यमीतितम् मया सह त्वया वाच्यमेतद्विष्णोश्च सन्निधौ स्तम्भान्तो वीक्षितो धात्रा तत्र साक्ष्यहमच्युत इत्युक्त्वा केतकम् तत्र प्रणनाम पुनः पुनः
असत्यमपि शस्तं स्यात् आपदीत्यनुशासनं समीक्ष्य तत्राच्युतमायतश्रमं प्रणष्टहर्षं तु ननर्थहर्षात् उवाच तैनं परमार्थमच्युतं षण्ढात्तवाद सविधिस्ततोच्युतं तम्भाग्रमेतत् समुदीक्षितं हरे तत्रैव साक्षी ननु केतकं त्विदं ततो वदत्तत्र हि केतकं मृषा तदेति तद्धातृवचस्तदन्तिके हरिष तत्सत्यमितीव चिन्तयं चकार तस्मै विधये नम स्वयं षोडशैरुपचारैश्च पूजयामात तं विधिं विधिं प्रहर्तुं षडमग्निलिङ्गतः स ईश्वरस्तत्र बभूव साकृतिः समुत्थितः स्वामि विलोकनात् पुनः प्रकम्पपाणिः परिगृह्य तत्पदम् आभ्यन्तहीन वपुषि त्वयि मोहबुद्ध्या भूयान् विमर्शम् इह नावति कामनोत्तः सत्त्वं प्रसीद करुणाकरकश्फलं नौ मृष्टं क्षमस्व विहितं भवतैव केल्या ईश्वर उवाच वत्स प्रसन्नोऽस्मि हरे यतस्त्वम् ईशत्वमिच्छन् अपि सत्यवाक्यम् ब्रूयात् ततस्ते भविता जनेषु साम्यम् मया सत्कृतिरप्यलप्सि इतः परम् ते पृथगात्मनश्च क्षेत्रप्रतिष्ठोत्सवपूजनम् च इति देवः पुरा प्रीतः सत्येन हरये परम् तदौ सुसाम्यमत्यष्टम् देवसङ्घे च पश्यति इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् सप्तमोऽध्यायः ओम् ओम् अथ अष्टमोऽध्यायः ब्रह्मोपरिशिवस्य अनुग्रहः तन्दिकेश्वर उवाच ततर्जाधौ महादेवः पुरुषम् कञ्चिदद्भुतम् भैरवाक्यम् भ्रुवोर्मध्यात् ब्रह्मदर्पजिघांसया स वै तदा तत्र पातम् पतिम् प्रणम्य शिवमङ्गने किम् कार्यम् करवाण्यत्र शीघ्रम् आज्ञापय प्रभो वत्सयोऽयम् विधिः साक्षा जगताम् आद्यदैवतम् नूनम् मर्चय खड्गम् स्वम् जिग्मेन जवसा परम् तवै गृहीत्वैककरेण केशम् तत्पञ्चमम् दृप्तमसत्यभाषिणम् छित्त्या शिरोह्यस्य निहन्तमुद्यतः प्रकम्पयन् खड्गमतिस्फुटम् करै पिता तवोत्सृष्ट विभूषणाम्बर रघुत्तरीयामलकेश संहतिः प्रवान्तरम्भेव लतेव चञ्चलः पपाद वै भैरव पादपङ्कजे तावद्विधिम् ताद दिदृक्षुरच्युतः कृपालुरस्मद् प्रतिपाद पल्लवम् निशिच्य बाष्पैरवदत्कृताञ्जलिर्यथा शिशुः स्वम् पितरम् कलाक्षरम् अच्युत उवाच त्वया प्रयत्तेन पुरा हि दत्तम् यदस्य पञ्चाननमीश चिह्नम् तस्मात् क्षमस्वाद्यमनुग्रहार्हम् कुरु प्रसादम् विधयेहमुष्मै इत्यर्चितोच्युतेनेशस्तुष्ट सुरगनाङ्गने निवर्तयामास तदा भैरवम् ब्रह्मदण्डदः अधाहदेव कितवम् विधिम् विगतकन्धरम् ब्रह्मन् त्वम् अर्हनाकाङ्क्षी शठेशत्वम् समाश्चितः अनाथस्ते सत्कृतिर्लोके भूयत्स्थानोत्सवादिकम् ब्रह्मोवाच स्वामिन् प्रसीदाद्य महाविभूते मन्ये वरम् मे शिरसः प्रमोक्षम् नमस्तुभ्यम् भगवते बन्धवे विश्वयोनये सहिष्णवे च दोषानाम् शम्भवे शैलधन्वने ईश्वर उवाच अराजभयमेतद्वै जगत्सर्वम् नशिष्यति ततस्त्वम् जहि दण्डार्हम् वः को लोकधुरम् शिशो वरम् ददामि ते तत्र गृहान् दुर्लभम् वरम् वैतानिकेषु गृह्येषु यज्ञेषु च भवान् गुरुः निष्फलस्वधृते यज्ञः साङ्गश्च सह दक्षिणः अदाहदेव कितवम् केतकम् कूटसाक्षिणम् रेरे केतकदुष्टस्त्वम् षढदूरमितो व्रज ममापि प्रेम ते पुष्पे मा भूत्पूजास्वितः परम् इत्युक्ते तत्र देवेन केतकम् देवजातयः सर्वा निवारयामासुस्तत्पार्श्वद् अन्यतस्तदा केतक उवाच नमस्ते नाथ मे जन्म निष्फलम् भवदाज्ञया सफलम् क्रियताम् तादक्षम्यता मम किल्बिषम् ज्ञानाज्ञानकृतम् पापम् नाशयत्येव ते स्मृतिः तादृशे त्वयि दृष्टे मे मिथ्या दोषः कुतो भवेत् तथास्तु तस्तु भगवान् केतकेन सभास्थले न मे त्वद्वारणम् योग्यम् सत्यवागहमीश्वरः मदीयास्त्वाम् धरिष्यन्ति जन्मते सफलम् ततः त्वम् वै विदानव्याजेन ममोपरि भविष्यति इत्यनुगृह्य भगवान् केतकम् विधिमाधवौ विरराजसभामध्ये सर्वदेवैरभिष्टुतः इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् अष्टमोऽध्यायः ॐ ॐ अथ नवमोऽध्यायः शिवस्यात्मनो महेश्वर अभिधानम् नन्दिकेश्वर उवाच तत्रान्तरे तौ च नाथम् प्रणम्य विधिमाधमौ बद्धाञ्जलिपुटौ तूष्णीम् तश्चतुर्दक्षवामगौ तत्र संस्थाप्य तौ देवम् सकुटुम्बम् वरासने पूजयामाथ दुःपूज्यम् पुण्यैः पुरुषवस्तुभिः
पौरुषं प्राकृतं वस्तु ज्ञेयं दीर्घाल्पकालिकं हारनूपुरकेयूर किरीट मणिकुण्डलैः यज्ञसूत्रोत्तरीय स्रक्षौम माल्याङ्गुलीयकैः पुष्पताम्बूलकर्पूरचन्दनागुरुलेपनैः धूपदीपसितच्छत्र व्यञ्जनध्वजचामरैः अन्यै दिव्योपहारैश्च वाङ्मनोदीतवैभवैः पतियोगैः पश्वलभ्यैस्तौ समार्चयतां पतिम् यद्यच्छ्रेष्ठतमं वस्तु पतियोग्यं हि तद्ध्वजः तद्वस्त्वखिलमीशोऽपि पारम्पर्यचिकीर्षया सभ्यानां प्रदतौ हृष्टः पृथक्तत्र यथाक्रमम् कोलाहलो महानासीत् तत्र तद्वस्तु गृह्णताम् तत्रैव ब्रह्मविष्णुभ्याम् चाचिदः शङ्करः पुरा प्रसन्नः प्राहतौ नम्रौ सस्मितम् भक्तिवर्धनः ईश्वर उवाच तुष्टोऽहम् अद्य वाम् वत्सौ पूजयास्मिन्महादिने दिनमे दत्ततः पुण्यम् भविष्यति महत्तरम् शिवरात्रिविख्यातातिथिरेषा मम प्रिया एतत्काले तु यः कुर्यात् पूजाम् मल्लिङ्गधेरयोः कुर्यात् जगतः कृत्यम् स्थितिसर्गादिकम् पुमान् शिवरात्रावहोरात्रम् निराहारोजितेन्द्रियः अर्चयेद् यो यथा न्यायम् यथा बलमवञ्चकः सफलम् मम पूजायाम् वर्षमेकम् निरन्तरम् तत्फलम् लभते सद्य शिवरात्रौ मदर्चनात् मद्धर्मवृद्धिकालोऽयम् चन्द्रकाल इवाम्बुधेः प्रतिष्ठाद्युत्सवो यत्र मामको मङ्गलायनः यत्पुनस्तम्भरूपेण स्वाविरासमहम् पुरा सकालो मार्गशीर्षेतु स्याद् आर्द्रारुक्ष अर्भकौ आर्द्राया मार्गशीर्षेतु यः पश्येन्मामुमासखम् तद्भैरमपि वालिङ्गम् स गुहादपि मे प्रियः अलम् दर्शनमात्रेण फलम् तस्मिन् दिने शुभे अभ्यर्चनम् चेदधिकम् फलम् वाचामगोचरम् रणरङ्ग तलेऽमुष्मिन् यदहम् लिङ्गवर्ष्मणा जृम्भितो लिङ्गवत्तस्मात् लिङ्गस्थानमिदम् भवेत् अनाद्यतमिदम् स्तम्भम् अनुमात्रम् भविष्यति तदर्शनार्थम् हि जगताम् पूजनार्थम् हि पुत्रकौ भोगावहमिदम् लिङ्गम् भुक्तिमुक्त्यैकसाधनम् दर्शनस्पर्शनध्यानाज्जन्तूनाम् जन्ममोचनम् अनलाचलसङ्गाचम् यदिदम् लिङ्गमुत्थितम् अरुणाचलमित्येव तदिदम् ख्यातिमेष्यति अत्र तीर्थम् च बहुधा भविष्यति महत्तरम् मुक्तिरप्यत्र जन्तूनाम् वासेन मरणेन च रथोत्सवादिकल्याणम् जनावासम् तु सर्वदः अत्र दत्तम् हुदम् जप्तम् सर्वम् कोटिगुणम् भवेत् मत्क्षेत्रादपि सर्वस्मात् क्षेत्रमेतन्महत्तरम् अत्र संस्मृतिमात्रेण मुक्तिर्भवति देहिनाम् तस्मान्महत्तरमिदम् क्षेत्रमत्यन्तशोभनम् सर्वकल्याणसम्पूर्णम् सर्वमुक्तिकरम् शुभम् अर्चयित्वात्र मामेव लिङ्गे लिङ्गिनमीश्वरम् सालोक्यम् चैव सामीप्यम् सारूप्यम् साष्टिरेव च सायुज्यमिति पञ्चयते क्रियादीनाम् फलम् मदम् सर्वेऽपि यूयम् सकलम् प्राप्स्यथाशु मनोरथम् नन्दिकेश्वर उवाच इत्यनुगृह्य भगवान् विनीतौ विधिमाधमौ यत्पूर्वम् प्रहतम् युद्धे तयोः सैन्यम् परस्परम् तदुत्तापयदत्यर्थम् स्वशक्त्यामृतधारया तयोर्मौढ्यम् च वैरम् च व्यपनेतुमुवाचतौ सकलम् निष्कलम् चेति स्वरूपद्वयमस्ति मे नान्यस्य कस्यचित्तस्मात् अन्यः सर्वोऽप्यनीश्वरः पुरस्तात् स्तम्भरूपेण पश्चादरूपेण चार्भकौ ब्रह्मत्वम् निष्कलत्वम् प्रोक्तम् ईशत्वम् सकलम् तथा द्वयम् ममैव संसिद्धम् न मदन्यस्य कस्यचित् तस्मादीशत्वमन्येषाम् युवयोरपि न क्वचित् तदज्ञानेन वा मृत्तम् ईशमानम् महाद्भुतम् तन्निराकर्तुम् अत्रैवम् उत्थितोऽहम् रणक्षितौ त्यजतम् मानमात्मीयम् मयीशम् कुरुतम् मतिम् मत्प्रसादेन लोकेषु सर्वोऽप्यर्थः प्रकाशते गुरूक्तिर्व्यञ्जकम् तत्र प्रमाणम् वा पुनः पुनः ब्रह्मतत्त्वमिदम् गूढम् भवत्प्रीत्या भणाम्यहम् अहमेव परम् ब्रह्म मत्स्वरूपम् कलाकलम् ब्रह्मत्वादीश्वरश्चाहम् कृत्यम् मेनुग्रहादिकम् बृहत्वाद्ब्रह्मणत्वाच ब्रह्माहम् ब्रह्म केशवौ समत्वाद्व्यापकत्वाच तथैवात्माहमर्भकौ अनात्मानः परे सर्वे जीवा एव न संशयः अनुग्रहाद्यम् सर्गात्तम् जगत्कृत्यम् च पञ्चकम् ईशत्वादेव मे नित्यम् न मदन्यस्य कस्यचित् आदौ ब्रह्मत्वबुद्ध्यर्थम् निष्कलम् लिङ्गमुत्थितम् तस्माद् अज्ञातमीशत्वम् व्यक्तम् द्योतयितुम् हि वाम् सकलोऽहमथो जातः साक्षाद् ईशस्तु तत्क्षणात् सकलत्वमथो ज्ञेयम् ईशत्वम् मयि सत्वरम् यदिदम् निष्कलम् स्तम्भम् मम ब्रह्मत्वबोधकम् लिङ्गलक्षणयुक्तत्वान् मम लिङ्गम् भवेदिदम् तदिदम् नित्यमभ्यर्च युवाभ्याम् अत्र पुत्रकौ मदात्मकमिदम् नित्यम् मम सान्निध्यकारणम्
महत्पूज्यमिदं नित्यम् अभेदाल्लिङ्गलिङ्गिनोः यत्र प्रतिष्ठितं येन मदीयं लिङ्गमीदृशं तत्र प्रतिष्ठितः सोऽहम् अप्रतिष्ठोऽपि वत्सकौ मत्साम्यमेकं लिङ्गस्य स्थापने फलमीरितं द्वितीये स्थापिते लिङ्गे मदैक्यं फलमेव हि लिङ्गं प्राधान्यतस्थाप्यं तथा भेरं तु गौणकं लिङ्गाभावेन तत्क्षेत्रं सर्वे सभेरम् अपि सर्वतः इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां नवमोऽध्यायः ॐ ॐ अथ दशमोऽध्यायः ब्रह्मविष्णुभ्यां पञ्चकृत्यमोङ्कारमन्त्रं चोपदिश्य शिवस्य अन्तर्धानं ब्रह्मविष्णूवूचतुः सर्गादिपञ्चकृत्यस्य लक्षणं ब्रूहि नो प्रभो शिव उवाच मत्कृत्यबोधनं गुह्यं कृपया प्रब्रवीमिमां सृष्टिस्थितिश्च संहारस्थिरोऽभावोऽप्यनुग्रहः पञ्चैव मे जगत्कृत्यं नित्यसिद्धमजाच्युतौ सर्गसंसारसम्ब्रह्मस्तत्प्रतिष्ठास्थितिर्मता संहारो मर्दनं तस्य तिरोभावस्तु दुःक्रमः तन्मोक्षो अनुग्रहस्तन्मे कृत्यमेवं हि पञ्चकं कृत्यमेतद् अवहत्यन्यत्तूष्णीं गोपुरबिम्बवत् सर्गादियच्चतुःकृत्यं संसारपरिजृम्भनं पञ्चमं मुक्तिहेतुर्वै नित्यं मयि च सुस्थिरं तदिदं पञ्चभूतेषु दृश्यते मामकैजनैः सृष्टिर्भूमौ स्थितिस्तोये संहारः पावके तथा तिरोभावे अनिले तद्वत् अनुग्रह इहाम्बरे सृज्यते धरया सर्वम् अद्भिः सर्वम् प्रवर्धते अर्ध्यते तेजसा सर्वम् वायुना चापनीयते व्योम्ना अनुगृह्यते सर्वम् येयम् एवम् हि सूरिभिः पञ्चकृत्यमिदम् वोढुम् ममास्ति मुखपङ्चकम् चतुर्दिक्षु चतुर्वक्त्रम् तन्मध्ये पञ्चमम् मुखम् युवाभ्याम् तपसा लब्धम् एतत्कृत्यद्वयम् सुतौ सृष्टिश्चित्यभिदम् भाग्यम् मत्तः प्रीतात् अतिप्रियम् तथा रुद्रमहेशाभ्याम् अन्यत्कृत्यद्वयम् परम् अनुग्रहाख्यम् केनापि लब्धुम् नैव हि शक्यते तत्सर्वम् पौर्विकम् कर्म युवाभ्याम् कालविस्मृतम् न तद्रुद्रमहेशाभ्याम् विस्मृतम् कर्म तादृशम् रूपे वेषे च कृत्ये च वाहने चासने दधा आयुधादौ च मत्साम्यम् अस्माभिस्तत्कृते कृतम् मध्याह्नविरहाद्वत्सौ मौढ्यम् वामेवमागतम् मज्ञाने सदिमैवम् स्यान्मानम् रूपम् महेशवत् तस्माद् मज्ञानसिद्ध्यर्थम् मन्त्रम् ओङ्कारनामकम् इतः परम् प्रजपतम् मामकम् मानभञ्जनम् उपादिशम् निजम् मन्त्रम् ओङ्कारम् गुरुमङ्गलम् ओङ्कारो मन्मुखाज्जज्ञे प्रथमम् मत्प्रबोधकः वाचकोऽयमहम् वाच्यो मन्त्रोऽयम् हि मदात्मकः तदनुस्मरणम् नित्यम् ममानुस्मरणम् भवेत् अकार उत्तरात् पूर्वम् उकारः पश्चिमाननात् मकारो दक्षिणमुखाद् बिन्दुः प्राङ्मुखतस्तथा नादो मध्यमुखादेवम् पञ्चधासौ विजृम्भितः एकीभूतः पुनस्तद्वद् ओमित्येकाक्षरो भवत् नामरूपात्मकम् सर्वम् वेद भूतकुलद्वयम् व्याप्तमेतेन मन्त्रेण शिवशक्त्योश्च बोधकः अस्मात् पञ्चाक्षरम् जज्ञे बोधकम् सकलस्य तत् अकारादिक्रमेणैव नकारादि यथाक्रमम् अस्मात् पञ्चाक्षराज्जाता मातृकाः पञ्चभेदः तस्माच्चिरश्च दुर्वक्त्रात् त्रिपाद्गायत्रिदेवधि वेदः सर्वस्ततो जज्ञे ततो वै मन्त्रकोटयः तत्तन्मन्त्रेण सत्सिद्धिः सर्वसिद्धिरितो भवेत् अनेन मन्त्रकन्देन भोगो मोक्षश्च सिद्ध्यति सकला मन्त्रराजानः साक्षाद्भोगप्रदा शुभाः नन्दिकेश्वर उवाच पुनस्तयोस्तत्र तिरःपटम् गुरुः प्रकल्प्य मन्त्रम् च समादिशत्परम् निधाय तच्छीर्ष्णीकराम्बुजम् शनैर् उदङ्मुखम् संस्थितयोः सहाम्बिकः त्रिरुच्चारयाग्रहीन्मन्त्रम् यत्र तन्त्रोक्ति यन्त्रतन्त्रोक्तिपूर्वकम् शिष्यौ च तौ दक्षिणायाम् आत्मानम् च समर्पयत् प्रबद्धास्तौ किरतौ ददन्तिके तमो चतुर्देववरम् जगद्गुरुम् ब्रह्माच्युतावूचतुः नमो निष्कलरूपाय नमो निष्कलतेजसे नमः सकलनाथाय नमस्ते सकलात्मने नमः प्रणव वाच्याय नमः प्रणवलिङ्गिने नमः सृष्ट्यादिकर्त्रे च नमः पञ्चमुखाय ते पञ्चब्रह्मस्वरूपाय पञ्चकृत्याय ते नमः आत्मने ब्रह्मणे तुभ्यम् अनन्तगुणशक्तये सकलाकलरूपाय शम्भवे गुरवे नमः इति स्तुत्वा गुरुम् पद्यै ब्रह्मविष्णु च नेमतुः ईश्वर उवाच वत्सकौ सर्वतत्त्वम् च कथितम् दर्शितम् च वाम् जपदम् प्रणवम् मन्त्रम् देवीधीष्टम् मदात्मकम् ज्ञानम् च सुस्थिरम् भाग्यम् सर्वम् भवति शाश्वतम्
आर्द्रायं च चतुर्दश्यां तज्जाप्यं त्वक्षयं भवेत् सूर्यगत्या महाद्रायां एकं कोटिगुणं भवेत् मृगशीर्षान्तिमो भागः पुनर्वस्वादिमस्तदा आर्द्रासमं सदा ज्ञेयं पूजा होमादितर्पणे दर्शनं तु प्रभाते च प्रातःसङ्गतकालयोः चतुर्दशी तथा ग्राह्या निशीतव्यापिनी भवेत् प्रदोषव्यापिनी चैव परयुक्ता प्रशस्यते लिङ्गं बेरं च मे तुल्यं यजतां लिङ्गमुत्तमम् तस्माल्लिङ्गं परं पूज्यं बेरादपि मुमुक्षुभिः लिङ्गमोङ्कारमन्त्रेण बेरं पञ्चाक्षरेण तु स्वयमेव हि सद्रव्यैः प्रतिष्ठाप्यं वरैरपि पूजयेत् उपचारैश्च तन्मत्पदं सुलभं भवेत् इति शास्य तथा शिष्यौ तत्रैवान्तर्हितः शिवः ओम् इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां दशमोऽध्यायः ओम् ओम् अथ एकादशोऽध्यायः शिवलिङ्गपूजनदानप्रकाराः ऋषयवूचुः कथम् लिङ्गम् प्रतिष्ठाप्यम् कथम् वा तस्य लक्षणम् कथम् वा तत्समभ्यर्च्यम् देशे काले च केन हि सूत उवाच युष्मदर्थम् प्रवक्ष्यामि बुध्यताम् अवधानतः अनुकूले शुभे काले पुण्ये तीर्थे तटे तथा यथेष्टम् लिङ्गमारोप्यम् यत्र स्यान्नित्यमर्चनम् पार्थिवेन तथाप्येनम् तैजसेन यथा रुचि कल्पलक्षणसंयुक्तम् लिङ्गम् पूजाफलम् लभेत् सर्वलक्षणसंयुक्तम् सद्यः पूजाफलप्रदम् चरे विधिष्यते सूक्ष्मम् स्थावरे स्थूलमेव हि सलक्षणम् सपीठम् च स्थापये शिवनिर्मितम् मण्डलम् चतुरस्रम् वा त्रिकोणमथवा तथा खट्वाङ्गवन् मध्यसूक्ष्मम् लिङ्गपीठम् महाफलम् प्रथमम् मृच्छिलादिभ्यो लिङ्गम् लोहादिभिः कृतम् येन लिङ्गम् तेन पीठम् स्थावरे हि विधिष्यते लिङ्गम् पीठम् चरेत्वेकम् लिङ्गम् बाणकृतम् विना लिङ्गप्रमाणम् कर्तॄणाम् द्वादशाङ्गुलमुत्तमम् न्यूनम् चेत् फलमल्पम् स्यादधिगम् नैव दुष्यते कर्तुरेकाङ्गुलन्यूनम् चरेऽपि च तथैव हि आदौ विमानम् शिल्पेन कार्यम् देवगणैर्युतम् तत्र गर्भगृहे रम्ये दृढे दर्पणसन्निधे भूषितेन वरत्ने च दिग्द्वारे च प्रधानके नीलम् रक्तम् च वैडूर्यम् श्यामम् मारकदम् ददा मुक्ता प्रवालगोमेद वज्राणि नवरत्नकम् मध्ये लिङ्गम् महद्रव्यम् निक्षिपेत् सह वैदिके सम्पूज्य लिङ्गम् सद्याद्यैः पञ्चस्थाने यथाक्रमम् अग्नौ च हुत्वा बहुधा हविषा शकुलम् च माम् अभ्यर्च्य गुरुमाचार्यमर्थैः कामैश्च बान्धवम् तद्याद्ऐश्वर्यमर्थिभ्यो जपम् अप्यजडम् तथा स्थावरम् जङ्गमम् जीवम् सर्वम् सन्तोषयत्ततः सुवर्णपूरिते श्वभ्रम् नवरत्नैश्च पूरिते सद्यादिब्रह्मचोच्चार्य ध्यात्वा देवम् परम् शुभम् उदीर्य च महामन्त्रम् ओङ्कारम् नादघोषितम् लिङ्गम् तत्र प्रतिष्ठाप्य लिङ्गम् पीठेन योजयेत् लिङ्गम् सपीठम् निक्षिप्य नित्यलेपेन बन्धयेत् एवम् बेरम् च संस्थाप्यम् तत्रैव परमम् शुभम् पञ्चाक्षरेण बेरम् तु उत्सवार्थम् बहिस्तथा बेरम् गुरुभ्यो गृह्णीया साधुभिः पूजितम् तु वा एवम् लिङ्गे च बेरे च पूजा शिवपदप्रदा पुनश्च द्विविधम् प्रोक्तम् स्थावरम् जङ्गमम् तथा स्थावरम् लिङ्गमित्याहुस्तरुगुल्मादिकम् तथा जङ्गमम् लिङ्गमित्याहु कृमिकीटादिकम् तथा स्थावरस्य च श्रूषा जङ्गमस्य च तर्पणम् तत्तत्सुखानुरागेण शिवपूजाम् विदुर्बुधाः पीठम् अम्बामयम् सर्वम् शिवलिङ्गम् च चिन्मयम् यथा देवी मुमामङ्गे धृत्वा तिष्ठति शङ्करः तथा लिङ्गमिदम् पीठम् धृत्वा तिष्ठति सन्ततम् एवम् स्थाप्य महालिङ्गम् पूजयेत् उपचारकैः नित्यपूजा यथाशक्ति ध्वजादिकरणम् तथा इति संस्थापयेल्लिङ्गम् साक्षात् शिवपदप्रदम् अथवा चरलिङ्गे तु षोडशैरुपचारकैः पूजये च यथान्यायम् क्रमा शिवपदप्रदम् आवाहनम् चासनम् च अर्घ्यम् पाद्यम् तथैव च तदङ्गाचमनम् चैव स्नानमभ्यङ्गपूर्वकम् वस्त्रम् गन्धम् तथा पुष्पम् धूपदीपनिवेदनम् नीराजनम् च ताम्बूलम् नमस्कारो विसर्जनम् अथवा अर्घ्यादिकम् कृत्वा नैवेद्यान्तम् यथाविधि अथाभिषेकम् नैवेद्यम् नमस्कारम् च तर्पणम् यथाशक्ति सदा कुर्यात् क्रमाशिवपदप्रदम् अथवा भानुषे लिङ्गे प्यार्षे दैवे स्वयम्भुवि स्थापिते अपूर्वके लिङ्गे सोपचारम् यथा तथा पूजोपकरणे दत्ते यत्किञ्चित् फलमश्नुते प्रदक्षिणा नमस्कारैः क्रमाशिवपदप्रदम् लिङ्गदर्शनमात्रम् वा नियमेन शिवप्रदम् मृत्पिष्टघोष
कृत्पुष्पैः करवीरेण वा फलैः गुडेन नवनीतेन भस्मनान्नैर्यथारुचिम् लिङ्गम् यत्तेन कृत्वान्ते यजेत् तदनुसारतः अङ्गुष्ठादावपि तथा पूजामिच्छन्ति केचन लिङ्गकर्मणि सर्वत्र निषेधोऽस्ति न कर्हिचित् सर्वत्र फलदाता हि प्रयासानुगुणम् शिवः अथवा लिङ्गदानम् वा लिङ्गमूल्यमथापि वा श्रद्धया शिवभक्ताय दत्तम् शिवपदप्रदम् अथवा प्रणवम् नित्यम् जपेत् दशसहस्रकम् सन्ध्ययोच सहस्रम् वा ज्ञेयम् शिवपदप्रदम् जपकाले मकारान्तम् मनःशुद्धिकरम् भवेत् समाधौ मानसम् प्रोक्तमुपांसु सार्वकालिकम् समानप्रवनम् चेदम् बिन्दुनादयुतम् विदुः अथ पञ्चाक्षरम् नित्यम् जपेत् अयुतमादरात् सन्ध्ययोच सहस्रम् वा ज्ञेयम् शिवपदप्रदम् प्रणवेनादिसंयुक्तम् ब्राह्मणानामिधिष्यते दीक्षायुक्तम् गुरोर्ग्राह्यम् मन्त्रम् ह्यदफलाप्तये कुम्भस्नानम् मन्त्रदीक्षा मातृकान्यासमेव च ब्राह्मणः सत्यभूतात्मा गुरुर्ज्ञानी विधिष्यते द्विजानाम् च नमः पूर्वम् अन्येषाम् च नमोऽन्तकम् स्त्रीणाम् च क्वचिदिच्छन्ति नमोऽन्ते च यथाविधि विप्रस्त्रीणा नमः पूर्वम् इदमिच्छन्ति केचन पञ्चकोटिजपम् कृत्वा सदाशिवसमो भवेत् एकद्वित्रिजधुक्कोट्या ब्रह्मादीनाम् पदम् व्रजेत् जपेत् अक्षरलक्षम् वा अक्षराणाम् हृदपृथक् अथवा अक्षरलक्षम् वा ज्ञेयम् शिवपदप्रदम् सहस्रम् तु सहस्राणाम् सहस्रेण दिनेन हि जपेन्मन्त्रादिष्टसिद्धिर्नित्यम् ब्राह्मणभोजनात् अष्टोत्तरसहस्रम् वै गायत्रीम् प्रातरेव हि ब्राह्मणस्तु जपेन्नित्यम् क्रमा शिवपदप्रदाम् वेदमन्त्राम् च सूक्तानि जपेन् नियममाश्रितः एकम् दशार्णमन्त्रम् च शतोनम् च तदूर्ध्वकम् अयुतम् च सहस्रम् च शतमेकम् विना भवेत् वेदपारायणम् चैव ज्ञेयम् शिवपदप्रदम् अन्यान् बहुतरान् मन्त्रान् जपेद् अक्षरलक्षतः एकाक्षराम् तथा मन्त्रान् जपेद् अक्षरकोटितः ततः परम् जपेत् चैव सहस्रम् भक्तिपूर्वकम् एवम् कुर्याद्यथा शक्ति क्रमा शिवपदम् लभेत् नित्यम् रुचिकरम् त्वेकम् मन्त्रमामरणान्तिकम् सहस्रम् ओमिति जपेत् सर्वाभीष्टम् शिवाज्ञया पुष्पारामादिकम् वापि तथा सम्मार्जनादिकम् शिवाय शिवकार्याते कृत्वा शिवपदम् लभेत् शिवक्षेत्रे तथा वासम् नित्यम् कुर्याच्च भक्तितः जडानामजडानाम् च सर्वेषाम् भुक्तिमुक्तिदम् तस्माद्वासम् शिवक्षेत्रे कुर्याद् आमरणम् बुधः लिङ्गाद्धस्तशतम् पुण्यम् क्षेत्रे मानुषके विदुः सहस्रारत्निमात्रम् तु पुण्यम् क्षेत्रे तथार्चके दैवलिङ्गे तथा ज्ञेयम् सहस्रारत्निमानदः धनुः प्रमाणसाहस्रम् पुण्यम् क्षेत्रे स्वयम्भुवि पुण्यक्षेत्रे सितावापि कूपाद्यम् पुष्कराणि च शिवगङ्गेति विज्ञेयम् शिवस्य वचनम् यथा तत्र स्नात्वा तथा दत्त्वा जपित्वा हि शिवम् व्रजेत् शिवक्षेत्रम् समाश्रित्य वसेद् आमरणम् तथा द्वाहम् दशाहम् मास्यम् वा तपिण्डीकरणम् तु वा आब्दिकम् वा शिवक्षेत्रे क्षेत्रे पिण्डमथापि वा सर्वपापविनिर्मुक्तः सद्य शिवपदम् लभेत् अथवा सप्तरात्रम् वा वसेद्वा पञ्चरात्रकम् त्रिरात्रमेकरात्रम् वा क्रमा शिवपदम् लभेत् वर्णानुगुणम् लोके स्वाचारात् प्राप्नुते नरः वर्णोद्धारेण भक्त्या च तत्फलातिशयम् नरः सर्वम् कृतम् कामनया सद्यः फलमवाप्नुयात् सर्वम् कृतमकामेन साक्षात् शिवपदप्रदम् प्रातर्मध्याह्नसायाह्नम् अहस्त्रिष्वेकदक्रमात् प्रातर्विधिकरम् ज्ञेयम् मध्याह्नम् कामिकम् तथा सायाह्नम् शान्तिकम् ज्ञेयम् रात्रावपि तथैव हि कालो निशीतो वै प्रोक्तो मध्ययामद्वयम् निशि शिवपूजाविशेषेण तत्काले अभीष्टसिद्धिदा एवम् ज्ञात्वा नरः कुर्वन् यथोक्तफलभाग् भवेत् कलौ युगे विशेषेण फलसिद्धिस्तु कर्मणा उक्तेन केनचिद्वापि ह्यधिकारविभेदः सद्वृत्तिः पापभीरुश्चेत् तत्तत्फलमवाप्नुयात् ऋषयवूचुः अथ क्षेत्राणि पुण्यानि समासात् कथयस्वनः सर्वा स्त्रियश्च वरुषा यान्याश्रित्य पदम् लभेत् सूतयोगिवरश्रेष्ठ शिवक्षेत्रागमांस्तथा सूत उवाच शृणुत श्रद्धया सर्वक्षेत्राणि च तदागमान् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् एकादशोऽध्यायः ओम् इति विरलियुम् ஸ்ரீ சிவமகாபுராணத்துல முதலாவது வித்யேஸ்வர சம்ஹிதையில பதினோரு அத்தியாயங்கள் பூர்த்தி பண்ணியிருக்கோம். அடுத்து
பன்னிரெண்டாவது அத்தியாயம் விதேசிதமிதையில ஆரம்பம். அது அடுத்து. ஓம் தத் சத். ஓம் வித்யேஸ்வர சம்ஹிதையில் போன செஷனில் 11வது அத்தியாயம் பூர்த்தியாச்சு. இப்போ 12வது அத்தியாயம் ஆரம்பிக்கும். ஓம் அதத்வாதசோத்யாயஹ சிவக்ஷேத்ர வர்ணனம். சூத உவாச சுணுத்வம் ரிஷயஃ ப்ராஜ்ஞா சிவக்ஷேத்ரம் விமுக்திதம் ததாகமாம் ததோ வக்ஷே லோக ரக்ஷார்த்தமேவஹி பஞ்சாஷத் கோடி விஸ்தீர்ணா சசைல வனகானனா சிவாக்ஞயா ஹி பிருத்திவீ லோகம் த்ருத்வா ச திஷ்டதி தத்ர தத்ர சிவக்ஷேத்ரம் தத்ர தத்ர நிவாசினாம் மோக்ஷார்த்தம் க்ருபயா தேவ க்ஷேத்ரம் கல்பிதவான் பிரபுஹு பரிக்ரஹாத்ருஷீணாம் ச தேவானாம் ச பரிக்ரஹாத் ஸ்வயம் பூதான்யதான்யானி லோக ரக்ஷார்த்தமேவ ஹி தீர்த்தே க்ஷேத்ரே சதா காரியம் ஸ்நான தான ஜபாதிகம் அந்யதா ரோக தாரித்ர்ய மூகத்வாத் யாப்னுயா நரஹ அதாஸ்மின் பாரதே வருஷே ப்ராப்னோதி மரணம் நரஹ ஸ்வயம் பூஸ்தான வாசேன புனர்மானுஷ்யமாப்னுயாத் க்ஷேத்ரே பாபஸ்ய கரணம் த்ருடம் பவதி பூசுராஹ புண்யக்ஷேத்ரே நிவாசேஹி பாபம் மண்வபி நாசரேத் ஏன கேனாபி உபாயேன புண்யக்ஷேத்ரே வசே நரஹ சிந்தோ சதநதீ தீரே சந்தி க்ஷேத்ரான்யநேகஜஹ சரஸ்வதீ நதீ புண்யா ப்ரோக்தா ஷஷ்டிமுகா ததா தத்தத்தீரே வசேத் ப்ராஜ்ஞக்ரமாத் ப்ரஹ்மபதம் லபேத் ஹிமவத்கிரிஜா கங்கா புண்யா சதமுகா நதீ தத்தீரே சைவ காஷ்யாதி புண்யக்ஷேத்ராண்யநேகஜஹ தத்ர தீரம் பிரசஸ்தம் ஹி மிருகே மிருக ப்ரஹஸ்பதௌ சோனபத்ரோ தசமுகஹ புண்யோ அபீஷ்டஃபலப்ரதஹ தத்ர ஸ்நானோபவாசேன பதம் வைநாயகம் லபேத் சதுர்விம்சமுகா புண்யா நர்மதா ச மகாநதீ தஸ்யாம் ஸ்நானேன வாசேன பதம் வைஷ்ணவமாப்னுயாத் தமசா த்வாதசமுகா ரேவா தசமுகா நதீ கோதாவரி மகாபுண்யா ப்ரஹ்மகோவதநாசினி ஏகவிம்சமுகா ப்ரோக்தா ருத்ரலோகப்ரதாயினி கிருஷ்ணாவேணி புண்ணியநதீ சர்வபாபக்ஷயாவஹா சாஷ்டாதசமுகா ப்ரோக்தா விஷ்ணுலோகப்ரதாயினி துங்கபத்ராதசமுகா ப்ரஹ்மலோகப்ரதாயினி சுவர்ணமுகரீ புண்ணியா ப்ரோக்தா நவமுகா ததா தத்ரேவ சுப்ரஜாயந்தே ப்ரஹ்மலோகச்சுதா ததா சரஸ்வதீ ச பம்பா ச கன்யா ஸ்வேதநதீ சுபா ஏதாசாம் தீரவாசேன இந்திரலோகமவாப்னுயாத் சஹ்யாத்ரிஜா மகாபுண்யா காவேரீதி மகாநதி சப்தவிம்சமுகா ப்ரோக்தா சர்வாபீஷ்டப்ரதாயினி தத்தீரா ஸ்வர்கதாஶ்சைவ ப்ரஹ்ம விஷ்ணு பதப்ரதாஹ சிவலோகப்ரதாஶ்சைவ ததாபீஷ்டஃபலப்ரதாஹ நைமிஷே பதரே ஸ்நாயான்மேஷகே ச குரௌரவௌ ப்ரஹ்மலோகப்ரதம் வித்யா ததஃ பூஜாதிகம் ததா சிந்து நத்யாம் ததா ஸ்நானம் சிம்ஹே கர்க்கடகேரவௌ கேதாரோதகபானம் ச ஸ்நானம் ச ஞானதம் விதுஹு கோதாவர்யாம் சிம்ஹமாசே ஸ்நாயா சிம்ஹ ப்ருஹஸ்பதௌ சிவலோகப்ரதமிதி சிவேனோக்தம் ததா புரா யமுனாசோனயோ ஸ்நாயாத் குரௌ கன்யாகதேரவௌ தர்மலோகே தந்திலோகே மகாபோகப்ரதம் விதுஹு காவேரியாம் ச ததா ஸ்நாயா துலாகேதூரவௌ குரௌ விஷ்ணோர்வச்சனமாஹாத்மியா சர்வாபீஷ்டப்ரதம் விதுஹு விருஷ்டிகே மாதி சம்ப்ராப்தே ததார்க்கே குரு விருஷ்டிகே நர்மதாயாம் நதீ ஸ்நானாத் விஷ்ணுலோகமவாப்னுயாத் சுவர்ணமுகரீ ஸ்நானம் சாபகே ச குரௌரவௌ சிவலோகப்ரதமிதி ப்ரஹ்மணோ வச்சனம் ததா சிவலோகப்ரதமிதி ப்ரஹ்மணோ வச்சனம் யதா மிருகமாசீத் ததா ஸ்நாயாத் ஜாஹ்னவ்யா மிருககே குரௌ சிவலோகப்ரதமிதி ப்ரஹ்மணோ வச்சனம் யதா ப்ரஹ்ம விஷ்ணோஃ பதே புக்த்வா ததந்தே ஜ்ஞானமாப்னுயாத் கங்காயாம் மாகமாசேது ததா கும்பகதே ரவௌ ஸ்ராத்தம் வா பிண்டதானம் வா திலோதகதம் திலோதகமதாபி வா வம்சத்வய பித்ருநாம் ச குலகோட்யுத்தரம் விதுஹு கிருஷ்ணாவேண்யாம் பிரசம்சந்தி மீனகே ச குரௌரவௌ தத்தத் தீர்த்தே ச தன்மாசீ ஸ்நானம் இந்திரபதப்ரதம் கங்காம் வா சஹ்யஜாம் வாபி சமாசிரித்ய வசே புதஃ தத்காலகிருத பாபஸ்ய க்ஷயோ பவதி நிச்சிதம் ருத்ரலோகப்ரதான்யேவ சந்தி க்ஷேத்ராண்யநேகஜஹ தாம்ரபர்ணீ வேகவதி ப்ரஹ்மலோகஃபலப்ரதே தயோஸ்தீரே ஹி சந்தியேன
क्षेत्राणि स्वर्गदानि च सन्ति क्षेत्राणि तन्मध्ये पुण्यदानि च भूरिचः तत्र तत्र वसन् प्राज्ञस्तादृशं च फलं लभेत् सदाचारेण सद्वृत्या सदा भावनयापि च वसे दयालुः प्राज्ञो वै नान्यथा तत्फलं लभेत् पुण्यक्षेत्रे कृतं पुण्यं बहुधा ऋद्धि मृच्छति पुण्यक्षेत्रे कृतं पापं महदन्वपि जायते तत्कालं जीवनार्थश्चेत् पुण्येन क्षयमेष्यति पुण्यमैश्वर्यदं प्राहुः कायिकं वाचिकं तथा मानसं च तथा पापं तादृशं नाशयेद्विजाः मानसं वज्रलेपं तु कल्पकल्पानुगं तथा ध्यानादेव हि सन्नश्येन्नान्यथा नाचमृच्छति वाचिकं जापजालेन कायिकं कायशोषणात् दानाधनकृतं नश्यन्नान्यथा कल्पकोटिभिः क्वचित् पापेन पुण्यं च वृद्धिपूर्वेण नश्यति बीजांशश्चैव वृद्ध्यंशो भोगांशः पुण्यपापयोः ज्ञाननाश्यो हि बीजांशो वृद्धिरुक्तप्रकारतः भोगांशो भोगनाश्यस्तु नान्यथा पुण्यकोटिभिः बीजप्ररोहे नष्टे तु शेषो भोगाय कल्पते देवाना पूजया चैव ब्राह्मणानां च दानतः ततोधिक्या च कालेन भोगः सद्यो भवेन्द्रणां तस्मात् पापम् अकृत्वैव वस्तव्यम् सुखमिच्छता इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां द्वादशोऽध्यायः ॐ ॐ अथ त्रयोदशोऽध्यायः सदाचारवर्णनम् ऋषयवूचुः सदाचारं श्रावयाशु येन लोकाञ्जयेर्बुधः धर्माधर्ममयान् ब्रूहि स्वर्गनारकदांस्तथा सूत उवाच सदाचारयुतो विद्वान् ब्राह्मणो नाम नामदः वेदाचारयुतो विप्रो हेतैरेकैकवान् द्विजः अल्पाचारोऽल्पवेदश्च क्षत्रियो राजसेवकः किञ्चिद् आचारवान् वैजः कृषिवाणिज्यकृत्तधा शूद्रब्राह्मण इत्युक्तः स्वयमेव हि कर्षकः असूयालुः परद्रोही चण्डालद्विजवुच्यते पृथिवीपालको राजा इतरे क्षत्रिया मताः धान्यादिक्रयवान् वैश्य इतरो वणिगुच्यते ब्रह्मक्षत्रियवैश्यानां शुश्रूषुः शूद्र उच्यते कर्षको वृषलो ज्ञेय इतरे चैव दस्यवः सर्वो ह्युषः प्राङ्मुखश्च चिन्तयेद्देवपूर्वकान् धर्मानर्थां च तत्क्लेशान् आयं च व्ययमेव च आयुर्द्वेषश्च मरणं पापं भाग्यं तथैव च व्याधिः पुष्टिस्तथा शक्तिः प्रातरुत्थानदिक्फलं दिशान्त्याम् दिशान्त्यया मोषा ज्ञेया यामार्घं सन्धिरुच्यते तत्काले तु समुत्थाय विन्मूत्रे विसृजेद्विजः गृहाद्दूरं ततो गत्वा बाह्यतः प्रावृतस्तथा उदङ्मुखः समाविश्य प्रतिबन्धेऽन्यदिङ्मुखः जलाग्निब्राह्मणादीनां देवानां नाभिमुख्यतः लिङ्गं पिधाय वामेन मुखं मन्येन पाणिनां मलमुत्सृज्य चोत्थाय तपश्येच्चैव तन्मलम् उद्धृतेन जलेनैव शौचं कुर्या जलाद्बहिः अथवा देवपितृर्षि तीर्थावतरणं विना सप्तं वा पञ्च वा तिस्रो गुदं संशोधयेन्मृदा लिङ्गे कर्कोटमात्रं तु गुदे प्रसर्विष्यते तदवुत्थाय शद्धस्तशौचं गण्डूषमष्टकं येन केन च पात्रेण काष्ठेन च जलाद्बहिः कार्यं सन्त्यज्य तर्जनीं दन्तधावनमीरितम् जलदेवा नमस्कृत्य मन्त्रेण स्नानमाचरेत् अशक्तः कण्ठदग्नं वा कटिदग्नमथापि वा आजानुजलमासिच्य मन्त्रस्नानं समाचरेत् देवादीं सर्पयेद्विद्वांस्तत्र तीर्थजलेन च धौतवस्त्रं समादाय पञ्चकच्छेन धारयेत् उत्तरीयं च किञ्चैव धार्यं सर्वेषु कर्मसु नद्यादितीर्थस्नाने तु स्नानवस्त्रं न शोधयेत् वापीकूपगृहादौ तु स्नानादूर्ध्वं नयेद्बुधः शिलादार्वादिकेवापि जले वापि स्थलेऽपि वा संशोध्य पीडयेद्वस्त्रं पितॄणां तृप्तये द्विजाः जाबालकोक्तमन्त्रेण भस्मना च त्रिपुण्ड्रकम् अन्यथा चेज्जले पापस्ततो नरकमृच्छति आपोहिष्टेति शिरसि प्रोक्षयेत् पापशान्तये यस्येति मन्त्रं पादे तु सन्धिप्रोक्षरमुच्यते पादे मूर्ध्नि हृदि चैव मूर्ध्नि हृत्पाद एव च हृत्पादमूर्ध्नि सम्प्रोक्ष्य मन्त्रस्नानं विदुर्बुधाः ईषत्स्पर्शे च दौ स्वास्थ्ये राजराष्ट्रभयेऽपि च अगत्यागतिकाले च मन्त्रस्नानं समाचरेत् प्रातः सूर्यानुवाकेन सायम् अग्न्यनुवाकतः
अपः पीत्वा तथा मध्ये पुनः प्रोक्षणमाचरेत् गायत्र्या जप मन्त्रान्ते त्रिरूर्ध्वम् प्राग् विनिक्षिपेत् मन्त्रेण तः चैकम् वै मध्ये अर्घ्यम् तु रवेर्द्विजाः अथ जाते च सायाह्ने भुवि पश्चिमदिङ्मुखः उद्धृत्य दद्यात् प्रातस्तु मध्याह्ने अङ्गुलिभिस्तथा अङ्गुलीनां च रन्ध्रेण जलम् लम्भम् पश्येदिवाकरम् आत्मप्रदक्षिणम् कृत्वा शुद्धा चमनमाचरेत् सायं मुहूर्तादर्वाक्तु कृता सन्ध्यावृथा भवेत् अकालात्काल इत्युक्तो दिनेऽतीते यथा क्रमम् दिवातीते च गायत्रीम् शतम् नित्यक्रमा जपेत् आदशाहात् परातीतम् गायत्रीम् लक्ष्यमभ्यसेत् मासातीते तु नित्ये हि पुनश्चोपनयम् चरेत् ईशो गौरी गुहो विष्णुर्ब्रह्मा चन्द्रश्च वै यमः एवम् रूपाम् च वै देवाम् तर्पयेत् अर्थसिद्धये ब्रह्मार्पणम् हृदः कृत्वा शुद्धा चमनमाचरेत् तीर्थदक्षिणधसृष्टे मठे मन्त्रालये बुधः तत्र देवालये वापि गृहे वा नियतस्थले सर्वान् देवा नमस्कृत्य स्थिरबुद्धिः स्थिरासनः प्रणवम् पूर्वमभ्यस्य गायत्रीमभ्यसे ततः जीवब्रह्मैक्यविषयम् बुद्ध्वा प्रणवमभ्यसेत् त्रैलोक्यसृष्टिकर्तारम् स्थितिकर्तारमच्युतम् संहर्तारम् तथा रुद्रम् स्वप्रकाशमुपास्महे ज्ञानकर्म कर्मेन्द्रियाणाम् च मनोवृत्तीन्द्रियस्तथा भोगमोक्षप्रदे धर्मे ज्ञाने च प्रेरयेत् सदा इत्थम् अर्थधियाध्यायन् ब्रह्म प्राप्नोति निश्चयम् इत्थम् अर्थधियाध्यायन् ब्रह्म प्राप्नोति निश्चयम् केवलम् वा जपे नित्यम् ब्राह्मण्यस्य च मूर्तये सहस्रमभ्यसेन्नित्यम् प्रातर्ब्राह्मणपुङ्गवः अन्येषाम् च यथाशक्ति मध्याह्ने च शतम् जपेत् सायम् द्विदशकम् ज्ञेयम् शिखाष्टकसमन्वितम् मूलाधारम् समारभ्य द्वादशाशंस्थितास्तथा विद्ये च ब्रह्मविष्णी च जीवात्मपरमेश्वरान् ब्रह्मबुद्ध्या तदैक्यम् च सोऽहम् भावनया जपेत् तानेव ब्रह्मरन्ध्रादौ कायाद्बाह्ये च भावयेत् महत्तत्त्वम् समारभ्य शरीरम् तु सहस्रकम् एकैकस्मा जपादेकम् अतिक्रम्य शनैः शनैः परस्मिन् योजयेज्जीवम् जपतत्त्वमुदाहृतम् शतद्विदशकम् देहम् शिखाष्टकसमन्वितम् मन्त्राणाम् जप एवम् हि जयमादिक्रमाद्विदुः जपमादिक्रमाद्विदुः सहस्रम् ब्रह्मदम् विद्यात् शतम् ऐन्द्रम् पदम् विदुः इतरत्वात्मरक्षार्थम् ब्रह्मयोनिषु जायते दिवाकरमुपस्थाय नित्यमित्थम् समाचरेत् लक्षद्वादशयुक्तस्तु पूर्णब्राह्मण ईरितः गायत्र्यालक्षहीनम् तु वेदकार्येण योजयेत् आसप्ततेऽस्तु नियमम् पश्चात्प्रव्राजनम् चरेत् प्रातर्द्वादशसाहस्रम् प्रव्राजी प्रणवम् जपेत् दिने दिने त्वतिक्रान्ते नित्यमेवम् क्रमा जपेत् मासादौ क्रमशोऽतीते सार्धलक्षजपेन हि अत ऊर्ध्वमतिक्रान्ते पुनः प्रैषम् समाचरेत् एवम् कृत्वा रोषशान्तिर् अन्यथा रौरवम् रजेत् धर्मार्थयो ततो यत्नम् कुर्यात् कामीन चेतरः ब्राह्मणो मुक्तिकामः स्यात् ब्रह्मज्ञानम् सदाभ्यसेत् धर्मादर्थोऽर्थतो भोगो भोगाद्वैराग्यसम्भवः धर्माजितार्थभोगेन वैराग्यम् उपजायते विपरीतार्थभोगेन राग एव प्रजायते धर्मश्च द्विविधः प्रोक्तो द्रव्यदेहद्वयेन च द्रव्यम् युज्यादिरूपम् स्यात् तीर्थस्नानादिदैहिकम् धर्मेण धनमाप्नोति तपसा दिव्यरूपता निष्कामशुद्धिमाप्नोति शुद्ध्या ज्ञानम् न संशयः कृतादौ हि तपस्लाघ्यम् द्रव्यधर्मकलौ युगे कृते ध्याना ज्ञानसिद्धिस्त्रेतायाम् तपसा तथा द्वापरे यजनाज्ञानम् प्रतिमा पूजया कलौ यादृशम् पुण्यपापम् वा तादृशम् फलमेव हि द्रव्यदेहाङ्गभेदेन न्यूनवृद्धिक्षयादिकम् अधर्मो हिंसिकारूपो धर्मस्तु सुखरूपकः अधर्मा दुःखमाप्नोति धर्माद्वै सुखमेधते विद्या दुर्वृत्तितो दुःखम् सुखम् विद्यासु वृत्तितः धर्मार्जनमधः कुर्यात् भोगमोक्षप्रसिद्धये तकुटुम्बस्य विप्रस्य चतुर्धनयुतस्य च शतवर्षस्य वृत्तिम् तु दद्यात् तद्ब्रह्मलोकदम् चान्द्रायणसहस्रम् तु ब्रह्मलोकप्रदम् विदुः सहस्रस्य कुटुम्बस्य प्रतिष्ठाम् क्षत्रियश्चरेत् इन्द्रलोकप्रदम् विद्यादयुतम् ब्रह्मलोकदम् याम् देवताम् पुरस्कृत्य दानमाचरते नरः तत्तल्लोकमवाप्नोति इति वेदविदो विदुः अर्थहीनः सदा कुर्यात् तपसामर्जनम् दधा तीर्था च तपसा प्राप्यम् सुखम् अक्षय्यमश्नुते अर्थार्जनमथो वक्ष्ये
ज्ञायतस्सु समाहितः कृतात् प्रतिग्रहात् चैव याजनाच्च विशुद्धतः अदैन्यात् अनतिक्लेशात् ब्राह्मणो धनमर्जयेत् क्षत्रियो बाहुवीर्येण कृषिगोरक्षणाद्विजः न्यायाजिदस्य वित्तस्य दानासिद्धिम् समश्नुते ज्ञानसिद्ध्या मोक्षसिद्धिः सर्वेषाम् गुरुवनुग्रहात् मोक्षास्वरूपसिद्धिः स्यात् परानन्दम् समश्नुते सत्सङ्गा सर्वमेतद्वै नराणाम् जायते द्विजाः धनधान्यादिकम् सर्वम् देयम् वै गृहमेधिनाम् यद्यत्काले वस्तु जातम् फलम् वा धान्यमेव च तत्तत्सर्वम् ब्राह्मणेभ्यो देयम् वै हिरमिच्छताम् जलम् चैव सदा देयम् अन्नम् क्षुद्ध्याधिशान्तये क्षेत्रम् धान्यम् तथात्मान्नम् अन्नमेव चतुर्विधम् यावत्कालम् यदन्नम् वै भुक्त्वा श्रवणमेधते तावत्कृतस्य पुण्यस्य त्वर्थम् धातुर्न संशयः ग्रहीता हि गृहीतस्य दानादै तपसा तथा पापसंशोधनम् कुर्यात् अन्यथा रौरवम् व्रजेत् आत्मवित्तम् त्रिधा कुर्यात् धर्मवृद्ध्यात्मभोगतः नित्यम् नैमित्तिकम् काम्यम् कर्म कुर्यात् धर्मतः वित्तस्य वर्धनम् कुर्यात् वृद्ध्यांशेन हि साधकः हितेन मितमेध्येन भोगम् भोगांशतश्चरेत् कृष्यर्जिते दशांशम् हि देयम् पापस्य शुद्धये क्षेत्रे न कुर्या धर्मादि अन्यथा रौरवम् व्रजेत् अथवा पापबुद्धिः स्यात् क्षयम् वा सत्यमेष्यति वृद्धिवाणिज्यके देयम् षडंशम् च विचक्षणैः शुद्धप्रतिग्रहे देयम् चतुर्थांशम् द्विजोत्तमैः अकस्मादुत्तितेऽर्थैः देयमर्धम् द्विजोत्तमैः असत्प्रतिग्रहे सर्वम् दुर्दानम् सागरे क्षिपेत् आहूयदानम् कर्तव्यम् आत्मभोगसमृद्धये पृष्टम् सर्वम् सदा देयम् आत्मशक्त्यनुसारतः जन्मान्तरेर्णीः स्यात् अदत्ते पृष्टवस्तुनि परेषाम् च तथा दोषम् न प्रशंसेद्विचक्षणः विद्वेषेन तथा ब्रह्मन् श्रुतम् दृष्टम् च नोवदेत् न वदेत् सर्वजन्तूनाम् हृदि रोषकरम् बुधः सन्ध्ययो अग्निकार्यम् च कुर्यात् ऐश्वर्यसिद्धये अशक्तस्त्वेककाले वा सूर्याग्री च यथाविधि तण्डुलम् धान्यमाज्यम् वा फलम् कन्दम् हविस्तथा स्थालीपाकम् तथा कुर्यात् यथाकालम् यथाविधि प्रधानहोममात्रम् वा हव्याभावे समाचरेत् नित्यसन्धानमित्युक्तम् तमजस्रम् विदर्बुधाः अथवा जपमात्रम् वा सूर्यवन्दनमेव च एवम् आत्माथिनः कुर्युरर्थार्थी च यथाविधि ब्रह्मयज्ञरता नित्यम् देवपूजारतास्तथा अग्निपूजा परा नित्यम् गुरुपूजारतास्तथा ब्राह्मणानाम् तृप्तिकराः सर्वे स्वर्गस्य भागिनः इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् त्रयोदशोऽध्यायः ॐ अथ चतुर्दशोऽध्यायः अग्नियज्ञादिवर्णनम् ऋषयवूचुः अग्नियज्ञम् देवयज्ञम् ब्रह्मयज्ञम् तथैव च गुरुपूजाम् ब्रह्मतृप्तिम् क्रमेण ब्रूहिणः प्रभो सूत उवाच अग्नौ जुहोदि यद्द्रव्यम् अग्नियज्ञस्य उच्यते ब्रह्मचर्याश्रमस्थानाम् समिधाधानने एव हि समिदग्नौ व्रताद्यम् च विशेष यजनादिकम् प्रथमाश्रमिणाम् एवम् यावद् औपासनम् द्विजाः आत्मन्यारोपिताग्नीनाम् वनिनाम् यतिनाम् द्विजाः इदम् च मितमेध्यानम् स्वकाले भोजनम् हुतिः औपासनाग्निसन्धानम् समारभ्य सुरक्षितम् कुण्डे वाप्यत भाण्डे वा तदजस्रम् समीरितम् अग्निमात्मन्यरण्याम् वा राजदैववशाध्रुवम् अग्नित्यागभयादुक्तम् समारोपितमुच्यते सम्पत्करी तथा ज्ञेया सायमग्न्याहुतिर्द्विजाः आयुष्करीति विज्ञेया प्रातः सूर्याहुतिस्तथा अग्नियज्ञो ह्यम् प्रोक्तो दिवा सूर्यनिवेचनात् इन्द्रादीन् सकलान् देवानुद्दिश्याग्नौ जुहोति यत् देवयज्ञम् हि तद्विद्या स्थालीपाकादिकान् क्रतून् चौलादिकम् तथा ज्ञेयम् लौकिकाग्नौ प्रतिष्ठितम् ब्रह्मयज्ञम् द्विजः कुर्यात् देवानाम् तृप्तये सकृत् ब्रह्मयज्ञ इति प्रोक्तो वेदस्य अध्ययनम् भवेत् नित्यानन्तरमासोऽयम् ततस्तु न विधीयते अनग्नौ देवयजनम् शृणुत श्रद्धयादराद् आदिसृष्टौ महादेवः सर्वज्ञः करुणाकरः सर्वलोकोपकारार्थम् वारान् कल्पितवान् प्रभुः संसारवैद्यः सर्वज्ञः सर्वभेषज भेषजम् आदावारोग्यदम् वारम् स्ववारम् कृतवान् प्रभुः
सम्पत्करं सुमायाया वारं च कृतवांस्ततः जनने दुर्गतिक्रान्ते कुमारस्य ततःपरम् आलस्य दुरितक्रान्ते वारं कल्पितवान् प्रभुः रक्षकस्य तथा विष्णोर्लोकानां हितकाम्यया पुष्ट्यर्थं चैव रक्षार्थं वारं कल्पितवान् प्रभुः आयुष्करं ततो वारम् आयुषां कर्तुरेव हि त्रैलोक्यसृष्टिकर्तुर्हि ब्रह्मणः परमेष्ठिरः जगदायुष्य सिद्ध्यर्थं वारं कल्पितवान् प्रभुः आदौ त्रैलोक्य वृद्ध्यर्थं पुण्यपापे प्रकल्पिते तयोः कर्त्रोस्तथो वारं इन्द्रस्य च यमस्य च भोगप्रदं मृत्युहरं लोकानां च प्रकल्पितम् आदित्यादीन् स्वस्वरूपान् सुखदुःखस्य सूचकान् वारे चान् कल्पयित्वादौ ज्योतिश्चक्रप्रतिष्ठितान् स्वस्ववारे तु तेषां तु पूजा स्वस्वफलप्रदा आरोग्यं सम्पदश्चैव व्याधीनां शान्तिरेव च पुष्टिरायुश्च तथा भोगो मृतेर्हानिर्यथाक्रमम् वारक्रमफलम् प्राहुर्देवप्रीतिपुरःसरम् अन्येषाम् अपि देवानाम् पूजायाः फलतः शिवः देवानाम् प्रीतये पूजा पञ्चधैव प्रकल्पिता तत्तन्मन्त्रजपो होमो दानम् चैव तपस्तथा स्थण्डिले प्रतिमायाम् च यज्ञौ ब्राह्मणविग्रहे समाराधनमित्येवम् षोडशैर् उपचारकैः उत्तरोत्तरवैशिष्ट्यात् पूर्वाभावे तथोत्तरम् नेत्रयो शिरसो रोगे तथा कुष्ठस्य शान्तये आदित्यम् पूजयित्वा तु ब्राह्मणान् भोजये ततः दिनम् मासम् तथा वर्षम् वर्षत्रयमथापि वा प्रारब्धम् प्रबलम् चेत्स्यान् नश्येद् रोगजरादिकम् जपाद्यमिष्टदेवस्य वारादीनाम् फलम् विदुः पापशान्तिर्विशेषेण ह्यादिवारो निवेदयेत् आदित्यस्यैव देवानाम् ब्राह्मणानाम् विशिष्टदम् सोमवारे च लक्ष्म्यादीन् सम्पदर्थम् यजेद्बुधः आज्यान्नेन तथा विप्रान् सपत्नीकाम् च भोजयेत् काल्यादीन् भौमवारे तु यजेत् रोगप्रशान्तये माशमुद्गाढकान्नेन ब्राह्मणाम् चैव भोजयेत् सौम्यवारे तथा विष्णुम् दध्यन्नेन यजेद्बुधः पुत्रमित्रकलत्रादि पुष्टिर्भवति सर्वदा आयुष्कामो गुरुवारे देवानाम् पुष्टिसिद्धये उपवीतेन वस्त्रेण क्षीराज्येन यजेद्बुधः भोगातम् भृगुवारे तु यजेद्देवान् समाहितः षड्रसोपेतमन्नम् च दद्याद्ब्राह्मणतृप्तये स्त्रीणाम् च तृप्तये तद्वद् देयम् वस्त्रादिकम् शुभम् अपमृत्युहरे मन्दे रुद्रादीम् च यजेद्बुधः तिलहोमेन दानेन तिलान्नेन च भोजयेत् इत्थम् यजम् च विबुधान् आरोग्यादिफलम् लभेत् देवानाम् नित्यजने विशेषयजनेऽपि च स्नाने दाने जपे होमे ब्राह्मणानाम् च दर्पणे तिथिनक्षत्रयोगे च तत्तद्देवप्रपूजने आदिवारादिवारेषु सर्वज्ञो जगदीश्वरः तद्दद्रूपेण सर्वेषाम् आरोग्यादिफलप्रदः देशकालमनुसारेण तथा पात्रानुसारदः द्रव्यम् श्रद्धानुसारेण तथा लोकानुसारदः तारतम्यक्रमादेव स्वारोग्यादीन् प्रयच्छति शुभादावशुभान्ते च जन्मर्क्षेषु गृहे गृही आरोग्यादिसमृद्ध्यर्थम् आदित्यादीन् ग्रहान् यजेत् तस्माद्वै देवयजनम् सर्वाभीष्टफलप्रदम् स मन्त्रकम् ब्राह्मणानाम् अन्येषाम् चैव तान्त्रिकम् यथाशक्त्यनुरूपेण कर्तव्यम् सर्वदा नरैः सप्तस्वपि च वारेषु नरैः शुभफलेप्सुभिः दरिद्रास्तपसा देवान् यजेद् आढ्योधनेन हि पुनश्चैवम् विधिम् धर्मम् कुरुते श्रद्धया सह पुनश्च भोगान् विविधान् भुक्त्वा भूमौ प्रजायते छायाम् जलाशयम् ब्रह्म प्रतिष्ठाम् धर्मसञ्चयम् सर्वम् च वित्तवान् कुर्यात् सदा भोगप्रसिद्धये कालाच्च पुण्यपाकेन ज्ञानसिद्धिः प्रजायते इमम् शृणुतेऽध्यायम् पठते वा नरो द्विजाः श्रवणस्योपकर्ता च देवयज्ञफलम् लभेत् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् चतुर्दशोऽध्यायः ॐ अथ पञ्चदशोऽध्यायः देवयज्ञादिषु देशकालपात्रादिवर्णनम् ऋषय ऊचुः देशादीन् क्रमशो ब्रूहि सूतः सर्वार्थवित्तम सूत उवाच शुद्धम् गृहम् समफलम् देवयज्ञादिकर्मसु ततो दशगुणम् गोष्ठम् जलतीरम् ततो दशगुणम् बिल्व तुलस्यश्वत्थमूलकम् ततो देवालयम् विद्यास्तीर्थतीरम् ततो दशगुणम् नद्यास्तीर्थनद्यास्ततो दश तप्त गङ्गानदीतीर्थम् तस्या
दशगुणं भवेत् गंगा गोदावरी चैव कावेरी ताम्रपर्णिका सिन्धुश्च सरयूरेव सप्तगङ्गाः प्रकीर्तिताः ततोऽभ्यतीरे दश च पर्वताग्रे ततो दशम् सर्वस्मादधिकं ज्ञेयं यत्र वा रोचते मनः कृते पूर्णफलं ज्ञेयं यज्ञदानादिकं तथा त्रेतायुगे त्रिपादं च द्वापरेऽर्धं सदा स्मृतं कलौ पादं तु विज्ञेयं तत्पादोनं ततोऽर्धके शुद्धात्मनः शुद्धदिनं पुण्यं समफलं विदुः तस्मादजगुणं ज्ञेयं रविसङ्क्रमणे बुधाः विषुवे तद्दजगुणम् अयने तद्दश स्मृतं तद्दश मृगसङ्क्रान्तौ तच्चन्द्रग्रहणे दश ततश्च सूर्यग्रहणे पूर्णं कालोत्तमे विदुः जगद्रूपस्य सूर्यस्य विषयोगाच रोगदम् अतस्तद्विषशान्त्यर्थं स्नानदानजपां चरेत् विषशान्त्यर्थकालत्वात् स कालः पुण्यतः स्मृतः जन्माक्षे च व्रतान्ते च सूर्यरागोपमं विदुः महतां सङ्गकालश्च कोट्यर्कग्रहणं विदुः तपोनिष्ठा ज्ञाननिष्ठा योगिनो यतयस्तथा पूजायाः पात्रमेते हि पापसंक्षयकारणम् चतुर्विंशतिलक्षं वा गायत्र्या जपसंयुतः ब्राह्मणस्तु भवेत्पात्रम् सम्पूर्णफलभोगदम् पतनात्रायत इति पात्रम् शास्त्रे प्रयुज्यते धातुश्च पातकात्राणात् पात्रमित्यभिधीयते गायकम् त्रायते पादात् गायत्रीत्युच्यते हि सा यथार्थहीनो लोकेऽस्मिन् परस्यार्थम् न यच्छति अथर्वान् इहयो लोके परस्यार्थं प्रयच्छति स्वयं शुद्धो हि पूतात्मा वरान् सन्त्रातुमर्हति गायत्री जप शुद्धो हि शुद्धब्राह्मणमुच्यते तस्माद्दाने जपे होमे पूजायां सर्वकर्मणि दानं कर्तुं तथा त्रातुं पात्रत्वं ब्राह्मणोऽर्हति अन्नस्य क्षुदितं पात्रं नारी नरमयात्मकं ब्राह्मणं श्रेष्ठमाहूय यत्कालेषु समाहितं तदर्थं शब्दमर्थं वा तद्बोधकमभीष्टदम् इच्छावतः प्रदानं च सम्पूर्णफलदं विदुः यत्प्रश्नानन्तरं दत्तं तदर्थफलदं विदुः यत्सेवकाय दत्तं स्यात् तत्पादफलदं विदुः जातिमात्रस्य विप्रस्य दीनवृत्ते द्विजर्षभाः दत्तमर्थं हि भोगाय भूर्लोके दशवार्षिकं वेदयुक्तस्य विप्रस्य स्वर्गे हि दशवार्षिकं गायत्रीजपयुक्तस्य सत्यं हि दशवार्षिकं विष्णुभक्तस्य विप्रस्य दत्तं वैकुण्ठदं विदुः शिवभक्तस्य विप्रस्य दत्तं कैलासदं विदुः तत्तल्लोकोपभोगार्थं सर्वेषां दानमिष्यते दशाङ्गमन्नं विप्रस्य भानुवारे ददन्नरः परजन्मनि चारोग्यं दशवर्षं समश्नुते बहुमानमधाह्वानम् अभ्यङ्गं पादसेवनं वासो गन्धाद्यर्चनं च घृतापूपरसोत्तरं षड्रसं व्यञ्जनं चैव ताम्बूलं दक्षिणोत्तरं गमश्चानुगमश्चैव स्वर्णदानं दशाङ्गकं दशाङ्गमन्नं विप्रेभ्यो दशम्यो वै ददन्नरः अर्कवारे तथारोग्यं शतवर्षं समश्नुते सोमवारादिवारेषु तत्तद्वारगुणे फलम् अन्नदानस्य विज्ञेयं भूर्लोके परजन्मनि सप्तस्वपि च वारेषु दशभ्यश्च दशाङ्गकम् अन्नं दत्त्वा शतं वर्षम् आरोग्यादिकमश्नुते एवं शतेभ्यो विप्रेभ्यो भानुवारे तदन्नरः सहस्रवर्षमारोग्यं सर्वलोके समश्नुते सहस्रेभ्य तथा दत्त्वा अयुतवर्षं समश्नुते एवं सोमादिवारेषु विज्ञेयं हि विपश्चिता भानुवारे सहस्राणां गायत्रीपूतचेतसाम् अन्नं दत्त्वा सत्यलोके यारोग्यादिसमश्नुते अयुतानां तथा दत्त्वा विष्णुलोके समश्नुते अन्नं दत्त्वा तु लक्षाणां रुद्रलोके समश्नुते बालानां ब्रह्मबुद्ध्या हि देयं विद्यार्थिभिर्नरैः यूनां च विष्णुबुद्ध्या हि पुत्रकामार्थिभिर्नरैः वृद्धानां रुद्रबुद्ध्या हि देयं ज्ञानार्थिभिर्नरैः बालस्त्रीभारतीबुद्ध्या बुद्धिकामै नरोत्तमैः लक्ष्मीबुद्ध्या युवस्त्रीषु भोगकामै नरोत्तमैः वृद्धासु पार्वतीबुद्ध्या देयम् आत्मार्थिभिर्जनैः शीलवृत्योञ्च वृत्त्या च गुरुदक्षिणयार्जितम् शुद्धद्रव्यम् इति प्राहुस्तत्पूर्णफलदं विदुः शुक्लप्रतिग्रहाद्दत्तं मध्यमं द्रव्यमुच्यते कृषिवाणिज्यकोपेतम् अधमं द्रव्यमुच्यते क्षत्रियाणां विषां चैव शौर्यवाणिज्यकार्जितम् उत्तमं द्रव्यमित्याहुः शुद्धा शूद्राणां भृतकार्जितम् स्त्रीणां धर्मार्तिनां द्रव्यं पैतृकं भर्तृकं तथा गवादीनां द्वादशानां चैत्रादिषु यथाक्रमम्
संभूय वा पुण्यकाले दद्यात् इष्टसमृद्धये गोभूतिलहिरण्याज्य वासो धान्यगुणानि च रौप्यं लवणकूष्माण्डं कन्याद्वादजकं तथा गोदानादत्तगव्येन गोमयेनोपकारिणां धनधान्याद्याश्रितानां दुरितानां निवारणं जलस्नेहाद्याश्रिघ्नानां दुरितानां तु गोजले कायिकादित्रयानां तु क्षीरदध्याज्यकैस्तथा तथा तेषां च पुष्टिश्च विज्ञेया हि विपश्चिता भूदानं तु प्रतिष्ठार्थम् इहश्चामुत्र च द्विजाः तिलदानं बलार्थं हि सदा मृत्युञ्जयं विदुः हिरण्यं जाठराग्नेस्तु वृद्धिदं वीर्यदं तथा आज्यं पुष्टिकरं विद्यात् वस्त्रम् आयुष्करं विदुः धान्यम् अन्नसमृद्ध्यर्थं मधुराहारदं गुडं रौप्यं रेतोभिवृद्ध्यर्थं षड्रसार्थं तु लावणं सर्वं सर्वसमृद्ध्यर्थं कूष्माण्डं पुष्टिदं विदुः प्राप्तिदं सर्वभोगानां यः चामुत्र च द्विजाः यावज्जीवनमुक्तं हि कन्यादानं तु भोगदम् पनसाम्रकपित्थानां वृक्षाणां फलमेव च कदल्याद्यौषधीनां च फलं गुल्मोद्भवं तथा माषादीनां च मुद्गानां फलं शाकादिकं तथा मरीचिर्सर्षपाद्यानां शाकोपकरणं तथा यदृतौ यत्फलं सिद्धं तद्देयं हि विपश्चिता श्रोत्रादीन्द्रियतृप्तिश्च सदा देया विपश्चिता शब्दादि दशभोगार्थं दिगादीनां च तुष्टिता वेदशास्त्रं समादाय बुद्ध्वा गुरुमुखात् स्वयं कर्मणां फलमस्तीति बुद्धिरास्तिक्यमुच्यते बन्धुराजभयाद्बुद्धिः श्रद्धा सा च कनीयसी सर्वाभावे दरिद्रस्तु वाचा वा कर्मणा यजेत् वाचिकं यजनं विद्यान् मन्त्रस्तोत्रजपादिकं तीर्थयात्राव्रतादिं हि कायिकं यजनं विदुः येन केनाप्युपायेन अल्पं वा यदि वा बहु देवतार्पणबुद्ध्या च कृतं भोगाय कल्पते तपश्चर्या च दानं च कर्तव्यम् उभयं सदा प्रतिश्रयं प्रदातव्यं स्ववर्णं गुणशोभितं देवानां तृप्तयेत्यर्थं सर्वभोगप्रदं बुधैः इहामुत्रोत्तमं जन्म सदा भोगं लभेत् बुधः ईश्वरार्पणबुद्ध्या हि कृत्वा मोक्षफलं लभेत् य इमं भटतेऽध्यायं य शृणोति सदा नरः तस्य वै धर्मबुद्धिश्च ज्ञानसिद्धिप्रजायते इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां पञ्चदशोऽध्यायः ॐ अथ षोडशोऽध्यायः पार्थिवपूजनप्रकारस्तत्फलानि च ऋषय ऊचुः पार्थिवप्रतिमापूजाविधानं ब्रूहि दत्तम् येन पूजाविधानेन सर्वाभीष्टमवाप्यते सूत उवाच सुसाधु पृष्टयुष्माभिः सदा सर्वार्थदायकम् सद्यो दुःखस्य शमनम् ऋणुत प्रभ्रवामवः अपमृत्युहरम् कालमृत्योश्चापि विनाशनम् सद्य कलत्र पुत्रादिधनधान्यप्रदम् द्विजाः अन्नादि भोज्यम् वस्त्रादि सर्वमुत्पद्यते यतः ततो मृदादिप्रतिमा पूजाभीष्टप्रदा भुवि पुरुषाणाम् च नारीणामधिकारोऽत्र निश्चितम् नद्याम् तडागे कूपे वा जलान्तम् मृदमाहरेत् संशोध्य गन्धचूर्णेन पेषयित्वा सुमुण्डपे हस्तेन प्रतिमां कुर्यात् क्षीरेण च सुसंस्कृताम् अङ्गप्रत्यङ्गकोपेताम् आयुधैः च समन्विताम् पद्मासनस्थिताम् कृत्वा पूजयेद् आदरेण हि विघ्नेशादित्यविष्णूनाम् अम्बायाश्च शिवस्य च शिवस्य शिवलिङ्गम् च सर्वदा पूजयेद्विदः षोडशैरुपचारैश्च कुर्यात्तत्फलसिद्धये पुष्पेण प्रोक्षणम् कुर्यात् अभिषेकम् समन्त्रकम् शाल्यन्नेनैव नैवेद्यम् सर्वम् कुडवमानतः गृहम् तु कुडवम् येयम् मानुषे प्रस्थमिष्यते दैवे प्रस्थत्रयम् योग्यम् स्वयम्भोः प्रस्थभञ्जकम् एवम् पूर्णफलम् विद्यात् अधिकम् वै द्वयम् त्रयम् सहस्रपूजया सत्यम् सत्यलोके लभे द्विजः द्वादशाङ्गुलमायामम् द्विगुणम् च ततोऽधिकम् प्रमाणम् अङ्गुलस्यैकम् तदूर्ध्वम् पञ्चकत्रयम् अयोदारुकृतम् पात्रम् शिवमित्युच्यते बुधैः तदष्टभागः प्रस्थः स्यात् तच्चतुष्कुडवम् मतम् दशप्रस्थम् शतप्रस्थम् सहस्रप्रस्थमेव च जलतैलादिगन्धानाम् यथा योग्यम् च मानदः मानुषाशस्वयम्भूनाम् महापूजेति कथ्यते अभिषेकादात्मशुद्धिर्गन्धात् पुण्यमवाप्यते आयुस्तृप्तिश्च नैवेद्यात् धूपात् अर्थम् अवाप्यते दीपाज्ञानमवाप्नोति ताम्बूलाद्भोगमाप्नुयात्
तस्मात् स्नानादिकं षट्कं प्रयत्नेन प्रसाधयेत् नमस्कारो जपश्चैव सर्वाभीष्टप्रदावुभौ पूजान्तेजसदा कार्यौ भोगमोक्षार्थिभिर्नरैः सम्पूज्य मनसा पूर्वं कुर्यात् तत्तत्सदा नरः देवानां पूजया चैव तत्तल्लोकमवाप्नुयात् तदवान्तरलोके च यथेष्टं भोग्यमाप्यते तद्विशेषान् प्रवक्ष्यामि शृणुत श्रद्धया द्विजाः विघ्नेश पूजया सम्यक् भूर्लोके अभीष्टमाप्नुयात् शुक्रवारे चतुर्थ्यां च सिते श्रावण भाद्रके भिषग्रक्षे धनुर्मासे विघ्नेशं विधिवद्यजेत् शतं पूजासहस्रं वा तत्सङ्ख्याकदिनैर्यजेत् देवाग्निश्रद्धया नित्यं पुत्रदं चेष्टदं नृणां सर्वपापप्रशमनं तत्तद्दुरितनाशनं वारपूजां शिवादीनाम् आत्मशुद्धिप्रदामिदुः तिथिनक्षत्रयोगानाम् आधारं सार्वकामिकं तथा वृद्धिक्षयाभावात् पूर्णब्रह्मात्मकं विदुः उदयादुदयं वारो ब्रह्मप्रभृतिकर्मणां तिथ्यादौ देवपूजा हि पूर्णभोगप्रदानृणां पूर्वभागपितॄणां तु इषियुक्तः प्रशस्यते परभागस्तु देवानां दिवायुक्तः प्रशस्यते उदयव्यापिनी ग्राह्य मध्याह्ने यदि सा तिथिः देवकार्ये तथा ग्राह्यास्तिथिरुक्षादिका शुभाः सम्यग् विचार्य वारादीन् कुर्यात् पूजा जपादिकं पूजार्यते अनेनेति वेदेष्वर्थस्य योजना पूर्वभोगफलसिद्धिश्च जायते तेन कर्मणां मनोभावां तथा ज्ञानम् इष्टभोगार्थयोजनात् पूजाशब्दार्थ एवं हि विसृतो लोकवेदयोः नित्यनैमित्तिकं कालात् सद्यः काम्ये स्पनुष्ठिते नित्यं मासं च पक्षं च वर्षं चैव यथाक्रमं तत्तत्कर्मफलप्राप्तिस्तादृक्पापक्षयक्रमात् महागणपतेः पूजा चतुर्थ्यां कृष्णपक्षके पक्षपापक्षयकरी पक्षभोगफलप्रदा चैत्रे चतुर्थ्यां पूजा च कृता मासफलप्रदा वर्षभोगप्रदा ज्ञेया कृता वै सिंहभाद्रके श्रावणादित्यवारे च सप्तम्यां हस्तभे दिने माघशुक्ले च सप्तम्याम् आदित्ययजनं चरेत् ज्येष्ठभाद्रकसौम्ये च द्वादश्यां श्रवणर्क्षके द्वादश्यां विष्णुयजनम् इष्टसम्पत्करं विदुः श्रावणे विष्णुयजनम् इष्टारोग्यप्रदं भवेत् गवादीन् द्वादशानर्थान् साङ्गान् दत्त्वात् यत्फलं तत्फलं समवाप्नोति द्वादश्यां विष्णुतर्पणात् द्वादश्यां द्वादशान् विप्रान् विष्णो द्वादशनामदः षोडशैरुपचारैश्च यजेत् तत्प्रीतिमाप्नुयात् एवं च सर्वदेवानां तत्तद्वादशनामकैः द्वादशब्रह्मयजनं तत्तत्प्रीतिकरं भवेत् कर्कटे सोमवारे च नवम्यां मृगशीर्षके अम्बां यजेद्भूतिकामः सर्वभोगफलप्रदाम् आश्वयुक् शुक्लनवमीं सर्वाभीष्टफलप्रदाम् आदिवारे चतुर्दश्यां कृष्णपक्षे विशेषतः आर्द्रायां च महार्द्रायां शिवपूजा विशिष्यते माघकृष्णचतुर्दश्यां सर्वाभीष्टफलप्रदा आयुष्करी मृत्युहरा सर्वसिद्धिकरी नृणां ज्येष्ठमासे महार्द्रायां चतुर्दशी दिनेऽपि च मार्गशीर्षार्द्रकायां वा षोडशैरुपचारकैः तत्तन्मूर्तिशिवं पूज्य तस्य वै पाददर्शनं शिवस्य यजनं येयं भोगमोक्षप्रदं नृणां वारादिदेव यजनं कार्तिके हि विशिष्यते कार्तिके मासि सम्प्राप्ते सर्वान् देवान्यजेद्बुधः दानेन तपसा होमैर्जपेन नियमेन च षोडशैरुपचारैश्च प्रतिमा विप्रमन्त्रकैः ब्राह्मणानां भोजनेन निष्कामार्तिकरो भवेत् कार्तिके देव यजनं सर्वभोगप्रदं भवेत् व्याधीनां हरणं चैव भवेद् भूतग्रहक्षयः कार्तिकादित्यवारेषु नृणाम् आदित्यपूजनात् तैलकार्षासदानात्तु भवेत् कुष्ठादिसंक्षयः हरीतकीमरीचीनां हरीतकीमरीचीनां वस्त्रक्षीरादिदानतः ब्रह्मप्रतिष्ठया चैव क्षयरोगक्षयो भवेत् दीप सर्षपदानाच्च अपस्मारक्षयो भवेत् कृत्तिका सोमवारेषु शिवस्य यजनं नृणां महादारिद्र्यशमनं सर्वसम्पत्करं भवेत् गृहक्षेत्रादिदाना च गृहोपस्करणादिना कृत्तिका भौमवारेषु स्कन्दस्य यजना नृणां दीपघण्टादिदानाद्वै वाक्सिद्धिरचिराद् भवेत् कृत्तिका सौम्यवारेषु विष्णोर्वै यजनं नृणां दध्योधनस्य दानं च स
तत्सन्तानकरं भवेत् कृत्तिका गुरुवारेषु ब्रह्मणो यजनाधनैः मधुस्वर्णाद्यदानेन भोगवृद्धिर्भवेन्द्रणां कृत्तिका शुक्रवारेषु गजगोमेडयाजनाद् गन्धपुष्पान्नदानेन भोग्यवृद्धिर्भवेन्द्रणां बन्ध्यासु पुत्रं लभते स्वर्णरौप्याभिधानतः कृत्तिकाशनिवारेषु दिक्पालानां च वन्दनं दिग्गजानां च नागानां सेतुपानां च पूजनम् त्रयम्बकस्य च रुद्रस्य विष्णोः पापहरस्य च ज्ञानदं ब्रह्मणश्चैव धन्वन्तर्यश्विनोस्तथा रोगापमृत्युहरणं तत्कालव्याधिशान्तिदम् लवणायासतैलानां माषादीनां च दानदः त्रिकटोफलगन्धानां जलादीनां च दानदः द्रवानां कवुनानां च प्रस्तेन फलमानतः स्वर्गप्राप्तिर्धनुर्मासे विषःकाले च पूजनम् शिवादीनां च सर्वेषां क्रमाद्वै सर्वसिद्धये शाल्यन्नस्य हविष्यस्य नैवेद्यं शस्तमुच्यते विधान्नस्य नैवेद्यं धनुर्मासे विशिष्यते मार्गशीर्षे अन्नदस्यैव सर्वम् इष्टफलम् भवेत् पापक्षयम् चेष्टसिद्धिम् चारोग्यम् धर्ममेव च सम्यग्वेद परिज्ञानम् तदनुष्ठानमेव च इहामुत्र महाभोगानन्दे योगम् च शाश्वतम् वेदान्तज्ञानसिद्धिम् च मार्गशीर्षान्नदो भवेत् मार्गशीर्षे शुषःकाले दिनत्रयमथापि वा यजेद्देवान् भोगकामो न धनुर्मासिको भवेत् यावत्सङ्गवकालम् तु धनुर्मासो विधीयते धनुर्मासे निराहारो मासमात्रम् जितेन्द्रियः आमध्यानम् जपेद्विप्रो गायत्रीम् वेदमातरम् पञ्चाक्षरादिकान् मन्त्रान् पश्चात् आसुप्तिकम् जपेत् ज्ञानम् लब्ध्वा च देहान्ते विप्रो मुक्तिमवाप्नुयात् अन्येषाम् नरनारीणाम् त्रिस्नानेन जपेन च सदा पञ्चाक्षरस्यैव विशुद्धम् ज्ञानमप्युत इष्टमन्त्रान् सदा जप्त्वा महापापक्षयम् लभेत् धनुर्मासे विशेषेण महानैवेद्यमाचरेत् शालितण्डुलभारेण मरीचप्रस्तकेन च गणनाद्वादशम् सर्वम् मध्वाजकुडवेन हि द्रोणयुक्तेन मुद्गेन द्वादश्यव्यञ्जनेन च द्वादशव्यञ्जनेन च घृतपक्वैरपूपैश्च मोदकैः शालिकादिभिः द्वादशैश्च दधिक्षीरै द्वादशप्रस्थकेन च नारिकेलफलादीनां तथा गणनया सह द्वादशक्रमुखैर्युक्तम् षत्त्रिंशत्पत्रकैर्युतम् कर्पूरखुरचूर्णेन पञ्चसौगन्धिकैर्युतम् ताम्बूलयुक्तम् तु यदा महानैवेद्यलक्षणम् महानैवेद्यमेतद्वै देवतार्पणपूर्वकम् वर्णानुक्रमपूर्वेण तद्भक्तेभ्यः प्रदापयेत् एवम् चौदननैवेद्याद्भूमौ राष्ट्रपतिर्भवेत् महानैवेद्यदानेन नरः स्वर्गमवाप्नुयात् महानैवेद्यदानेन सहस्रेण द्विजर्षभाः सत्यलोकम् च तल्लोके पूर्णमायुरवाप्नुयात् सहस्राणाम् च त्रिंशत्या महानैवेद्यदानतः तदूर्ध्वलोकमाप्यैव न पुनर्जन्मभाग्भवेत् सहस्राणाम् च षत्त्रिंशज्जन्म नैवेद्यमीरितम् तावन्नैवेद्यदानम् तु महापूर्णम् तदुच्यते महापूर्णस्य नैवेद्यम् जन्म नैवेद्यमिष्यते जन्म नैवेद्यदानेन पुनर्जन्म न विद्यते ऊर्जे मासीदिने पुण्ये जन्म नैवेद्यमाचरेत् सङ्क्रान्तिपादजन्मर्क्ष पौर्णमास्यादिसंयुते अब्दजन्मदिने कुर्यात् जन्म नैवेद्यमुत्तमम् मासान्तरेषु जन्मर्क्ष पूर्णयोगदिनेऽपि च मेलने च शनैर्वापि तावत्साहस्रमाचरेत् जन्म नैवेद्यदानेन जन्मार्पणफलम् लभेत् जन्मार्पणा शिवः प्रीतः स्वसायुज्यम् ददातिः इदम् सज्जन्म नैवेद्यम् शिवस्यैव प्रदापयेत् योनिलिङ्गस्वरूपेण शिवो जन्मनिरूपकः तस्माजन्मनिवृत्त्यर्थम् जन्मपूजा शिवस्य हि बिन्दुनादात्मकम् सर्वम् जगत्स्थावरजङ्गमम् बिन्दुःशक्ति शिवो नादः शिवशक्त्यात्मकम् जगत् नादाधारमिदम् बिन्दु बिन्द्वाधारमिदम् जगत् जगदाधारम् भूतौ तु बिन्दुनादो व्यवस्थितौ बिन्दुनादयुतम् सर्वम् सकलीकरणम् भवेत् सकलीकरणाज्जन्म जगत्प्राप्नोत्यदंशकम् बिन्दुनादात्मकम् लिङ्गम् जगत्कारणमुच्यते बिन्दुर्देवी शिवो नादः शिवलिङ्गम् तु कथ्यते तस्माजन्मनिवृत्त्यर्थम् शिवलिङ्गम् प्रपूजयेत् माता देवी बिन्दुरूपा नादरूपः शिवः पिता
पूजिताभ्यां पितृभ्यां तु परमानंद एव हि परमानंदलाभार्थं शिवलिंगं प्रपूजयेत्। सा देवी जगतां माता सशिवो जगतः पिता पित्रो शुश्रूषके नित्यं कृपाधिक्यं हि वर्धते। कृपयान्तर्गतैश्वर्यं पूजकस्य ददाति तस्मात् अन्तर्गतानन्दलाभार्थं मुनिपुङ्गवाः पितृमातृस्वरूपेण शिवलिङ्गं प्रपूजयेत्। भर्गः पुरुषरूपीः भर्गा प्रकृतिरुच्यते। अव्यक्तान्तरभीष्टानं गर्भः पुरुष उच्यते। सुव्यक्तान्तरभीष्टानं गर्भः प्रकृतिरुच्यते। पुरुषस्वादिगर्भो हि गर्भवाञ्जनको यतः पुरुषात् प्रकृतौ युक्तं प्रथमं जन्म कथ्यते। प्रकृतेर्व्यक्ततां यातं द्वितीयं जन्म कथ्यते। जन्म जन्तुर्मृत्युजन्म पुरुषात् प्रतिपद्यते। अन्यतो भाव्यते अवश्यं मायया जन्म कथ्यते। जीर्यते जन्मकालाद् यस्तस्माद् जीव इति स्मृतः। जन्यते तन्यते पाशैः जीवशब्दार्थ एव हि जन्मपाचनवृत्त्यर्थं जन्मलिङ्गं प्रपूजयेत्। भं वृद्धि गच्छतीत्यर्थात् भगः प्रकृतिरुच्यते। प्राकृते शब्दमात्राद्यैः प्राकृतेन्द्रियभोजनात् भगस्य दं भोगविधि शब्दार्थो मुख्यतः श्रुतः। मुख्यो भगस्तु प्रकृतिर्भगवान् शिव उच्यते। भगवान् भोगदाता हि नान्यो भोगप्रदायकः भगस्वामी च भगवान्। भर्ग इत्युच्यते बुधैः भगेन सहितं लिङ्गं भगं लिङ्गेन संयुतं। इहामुत्र च भोगार्थं नित्यभोगार्थमेव च भगवन्तं महादेवं शिवलिङ्गं प्रपूजयेत्। लोकप्रसविता सूर्यस्तच्चिह्नं प्रसवाद्भवेत्। लिङ्गे प्रसूतिकर्तारं लिङ्गिनं पुरुषो यजेत्। लिङ्गाथ लिङ्गार्थगमकं चिह्नं लिङ्गमित्यभिधीयते। लिङ्गमर्थं हि पुरुषं शिवं गमयतीत्यतः शिवशक्त्योश्च चिह्नस्य मेलनं लिङ्गमुच्यते। स्वचिह्नपूजनात् प्रीतश्चिह्नकार्यं न वीयते। चिह्नकार्यं तु जन्मादिं जन्माद्यं विनिवर्तते। प्राकृतैः पुरुषैश्चापि बाह्यान्तरसम्भवैः षोडशैरुपचारैश्च शिवलिङ्गं प्रपूजयेत्। एवमादित्यवारे हि पूजा जन्मनिवर्तिका। आदिवारे महालिङ्गं प्रणवेनैव पूजयेत्। आदिवारे पञ्चगव्यैर् अभिषेको विशिष्यते। गोमयं गोजलं क्षीरं दध्याद्यं पञ्चगव्यकं क्षीराद्यं च पृथक् चैव मधुना चेक्षुसारकैः। गव्यक्षीरान्ननैवेद्यं प्रणवेनैव कारयेत्। प्रणवं ध्वनिलिङ्गं तु नादलिङ्गं स्वयंभुवः। बिन्दुलिङ्गं तु यन्त्रं स्यान् मकारं तु प्रतिष्ठितम्। उकारं चरलिङ्गं स्यात् अकारं गुरुविग्रहम्। षड्लिङ्गपूजया नित्यं जीवन्मुक्तो न संशयः। शिवस्य भक्त्या पूजा हि जन्ममुक्तिकरी नृणां। रुद्राक्षधारणात् पादम् अर्धं वै भूतिधारणात् त्रिपादं मन्त्रजाप्या च पूजया पूर्णभक्तिमान् शिवलिङ्गं च भक्तं च पूज्य मोक्षं लभे नरः। य इमं भटतेऽध्यायं शृणुयाद्वा समाहितः तस्यैव शिवभक्तिश्च वर्धते सुदृढा द्विजाः। इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां षोडशोऽध्यायः। ॐ ॐ अथ सप्तदशोऽध्यायः। प्रणवपञ्चाक्षरमन्त्रमाहात्म्यं ऋषय ऊचुः। प्रणवस्य च माहात्म्यं षड्लिङ्गस्य महामुने शिवभक्तस्य पूजां च क्रमशो ब्रूहि नः प्रभो। सूत उवाच तपोधनैर्भवद्भिश्च सम्यक् प्रश्नस्त्वयं कृतः। अस्योत्तरं महादेवो जानाति स्म न चापरः। अथापि वक्ष्येतमहं शिवस्य कृपयैव हि शिवोऽस्माकं च युष्माकं रक्षां गृह्णात् भूरिजः। प्रोहि प्रकृतिजातस्य संसारस्य महोदधेः नवं नावान्वरमिति प्रणवं वै विदुर्बुधाः। प्रपञ्चो न नास्ति वो युष्माकं प्रणवं विदुः। प्रकर्षेण न येद्यस्मान्मोक्षं वः प्रणवं विदुः। प्रजापकानां योगिनां स्वमन्त्रपूजकस्य च सर्वकर्मक्षयं कृत्वा दिव्यज्ञानं तु नूतनं तमेव मायारहितं नूतनं परिचक्षते। प्रकर्षेण महात्मानं नवं शुद्धस्वरूपकं नूतनं वै करोतीति प्रणवं तं विदुर्बुधाः। प्रणवं द्विविधं प्रोक्तं सूक्ष्मस्थूलविभेदः। सूक्ष्मम् एकाक्षरं विद्या स्थूलं पञ्चाक्षरं विदुः। सूक्ष्मम् अव्यक्तपञ्चार्णं सुव्यक्तार्णं तथेतरं। जीवन्मुक्तस्य सूक्ष्मं हि सर्वसारं हि तस्य हि मन्त्रेणार्थानुसन्धानं स्वदेह विलयावधि स्वदेहे गलिते पूर्णं शिवं प्राप्नोति निश्चयः।
केवलं मंत्र जापीतु योगं प्राप्नोति निश्चयः शत्रिंशत् कोटि जापीतु निश्चयं योगमाप्नुयात् सूक्ष्मं च द्विविधं ज्ञेयं ह्रस्व दीर्घ विभेदतः अकारश्च उकारश्च मकारश्च ततः परं बिन्दुनादयुतं तद्धि शब्दकालकलान्वितं दीर्घप्रणवमेवं हि योगिनाम् एव हृद्गतं मकारं तन्त्रितत्वं हि ह्रस्व प्रणव उच्यते शिवशक्तिस्तयोरैक्यं मकारं तु त्रिकात्मकं ह्रस्वमेव हि जाप्यं स्यात् सर्वपापक्षयैषिणां भूवायु कनकार्णौद्योः शब्दाद्या च तथा दश आशान्वये दश पुनः प्रवृत्ता इति कथ्यते ह्रस्वमेव प्रवृत्तानां निवृत्तानां तु दीर्घकं व्याहृत्यादौ च मन्त्रादौ कामं शब्दकलायुतं वेदादौ च प्रयोज्यं स्यात् बन्धने सन्ध्ययोरपि नवकोटि च पाञ्जप्त्वा संशुद्धः पुरुषो भवेत् पुनश्च नवकोट्या तु पृथिवी जयमाप्नुयात् पुनश्च नवकोट्या तु यपां जयमवाप्नुयात् पुनश्च नवकोट्या तु तेजसां जयमाप्नुयात् पुनश्च नवकोट्या तु वायोर्जयमवाप्नुयात् आकाशजयमाप्नोति नवकोटिजपेन वै गन्धादीनां क्रमेणैव नवकोटिजपेन वै अहंकारस्य च पुनर्नवकोटिजपेन वै सहस्रमन्त्रजप्तेन नित्यशुद्धो भवेत् पुमान् ततः परं सुसिद्ध्यर्थं जपो भवति हि द्विजाः एवमष्टोदशतकोटिजप्तेन वै पुनः प्रणवेन प्रबुद्धस्तु शुद्धयोगमवाप्नुयात् शुद्धयोगेन संयुक्तो जीवन्मुक्तो न संशयः सदा जपन् सदा ध्यायन् शिवं प्रणवरूपिणं समाधिस्थो महायोगी शिव एव न संशयः ऋषिच्छन्दो देवदादीन्यस्य देहे पुनर्जपेत् प्रणवं मातृकायुक्तं देहेऽन्यस्य ऋषिर्भवेत् दशमातृषडध्वादि सर्वं न्यासफलं लभेत् प्रवृत्तानां च मिश्रानां स्थूलप्रणवमीष्यते क्रियातपोजपैर्युक्ता त्रिविधाः शिवयोगिनः धनादिविभवैश्चैव कराव्यङ्गैर्नमाधिभिः क्रियया पूजया युक्तः क्रियायोगीति कथ्यते पूजायुक्तश्च मितभुक् बाह्येन्द्रियजयान्वितः परद्रोहादिरहितस्तपो योगीति कथ्यते एतैर्युक्तः सदा शुद्धः सर्वकामादिवर्जितः सदा जपपरः शान्तो जपयोगीति तं विदुः उपचारे षोडशभिः पूजया शिवयोगिनाम् सालोक्यादिक्रमेणैव शुद्धो मुक्तिं लभे नरः जपयोगामथो वक्ष्ये जपयोगमथो वक्ष्ये गदतः शृणुत द्विजाः तपः कर्तुर्जपः प्रोक्तो यज्जपन् परिमार्ज्यते शिवनाम नमः पूर्वं चतुर्थ्यां पञ्चतत्त्वकं स्थूलप्रणवरूपं हि शिवपञ्चाक्षरं द्विजाः पञ्चाक्षरजपेनैव सर्वसिद्धिं लभे नरः प्रणवेनादिसंयुक्तं सदा पञ्चाक्षरं जपेत् गुरूपदेशं सङ्गम्य सुखवासेषु भूतले पूर्वपक्षे समारभ्य कृष्णभूतावधिद्विजाः माघं भाद्रं विशिष्टं तु सर्वकालोत्तमोत्तमम् एकवारं मिताशीतु वाग्यतो निर्यतेन्द्रियः स्वस्य राजपितॄणां च शुश्रूषणं च नित्यशः सहस्रजपमात्रेण भवेत् शुद्धोऽन्यथारुणीं पञ्चाक्षरं पञ्चलक्षं जपेत् शिवमनुस्मरन् पद्मासनस्थं शिवदं गङ्गाचन्द्रकलान्वितं वामोरुत्थितशक्त्या च विराजन्तं महागणैः मृगटङ्गधरं देवं वरदाभयपाणिकं सदानुग्रहकर्तारं सदाशिवमनुस्मरन् सम्पूज्य मनसा पूर्वं हृदि वा सूर्यमण्डले जपेत् पञ्चाक्षरीं विद्यां प्राङ्मुखशुद्धकर्मकृत् प्रातःकृष्णचतुर्दश्यां नित्यकर्मसमाप्य च मनोरमेषु चौदेशे नियतः शुद्धमानदः पञ्चाक्षरस्य मन्त्रस्य सहस्रं द्वादशं जपेत् वरये च स पत्नीकान् शैवान् वै ब्राह्मणोत्तमान् एकं गुरुवरं शिष्टं वरयेत् साम्बमूर्तिकम् ईशानं चाधपुरुषम् अघोरं वाममेव च सद्यो जातं च पञ्चैव शिवभक्तान् द्विजोत्तमान् पूजाद्रव्याणि सम्पाद्य शिवपूजां समारभेत् शिवपूजां च विधिवत् कृत्वा होमं समारभेत् मुखान्तं च सुसूत्रेण कृत्वा होमं समाचरेत् दशैकं वा शतैकं वा सहस्रैकमथापि वा कापिलेन घृतेनैव जुहुयात् स्वयमेव हि कारये शिवभक्तैर्वाप्यष्टोत्तरशतं बुधः होमान्ते दक्षिणादेया गुरोर्गोमिथुनं तथा ईशानादिस्वरूपांस्तान् गुरुं साम्बं विभाव्य च तेषां तत्सिक्तितो येन स्वशिरः स्नानमाचरेत् शत्रिंशत्कोटितीर्थेषु सद्य स्नानफलं लभेत् दशाङ्गमन्नं तेषां वै दद्याद्वै भक्तिपूर्वकम् पराबुद्ध्या गुरोः पत्नीम् ईशानादिक्रमेण तु
परमान्नेन सम्पूज्य यथा विभव विस्तरम् रुद्राक्ष वस्त्र पूर्वं च वटकापूपकैर्युतम् बलिदानं दधकृत्वा भूरी भोजनमाचरेत् ततः सम्प्राति देवेशं जपं तावत् समापयेत् पुरश्चरणमेवं तु कृत्वा मन्त्री भवेन्नरः पुनश्च पञ्चलक्षेण सर्वपापक्षयो भवेत् अतलादिसमारभ्य सत्यलोकावधिक्रमात् पञ्चलक्षजपात्तल्लोकैश्वर्यमवाप्नुयात् मध्ये मृतश्चेद् भोगान्ते भूमौ तज्जापको भवेत् पुनश्च पञ्चलक्षेण ब्रह्मसामीप्यमाप्नुयात् पुनश्च पञ्चलक्षेण सारूप्यैश्वर्यमाप्नुयात् आहत्य शतलक्षेण साक्षात् ब्रह्मतमो भवेत् कार्यब्रह्मण एवं हि सायुज्यं प्रतिपद्य वै यथेष्टं भोगमाप्नोति तद्ब्रह्म प्रलयावधि पुनः कल्पान्तरे वृत्ते ब्रह्मपुत्रस्य जायते पुनश्च तपसा दीप्तक्रमान्मुक्तो भविष्यति पृथ्व्यादिकार्यभूतेभ्यो लोका वै निर्मिताः क्रमात् पातालादि च सत्यान्तं ब्रह्मलोका चतुर्दश सत्यादूर्ध्वं क्षमान्तं वै विष्णुलोका चतुर्दश क्षमालोके कार्यविष्णुर्वैकुण्ठे वरपत्तने कार्यलक्ष्म्या महाभोगी रक्षां कृत्वा अभितिष्ठति तदूर्ध्वगा च शून्यन्तां लोकाष्टाविंशति स्थिताः शुचौ लोके तु कैलासे रुद्रो वै भूतहृत्स्थितः षडुत्तरा च पञ्चाशत् अहिंसां ता सुदुर्धकाः अहिंसा लोकमास्ताय ज्ञानकैलासके पुरे कार्यश्वरस्तिमिरोभावं सर्वान् कृत्वाभितिष्ठति तदन्ते कालचक्रं हि कालातीतस्ततः परम् शिवेनाभिष्टितस्तत्र कालश्चक्रेश्वराह्वयः माहिषद्धर्ममास्ताय सर्वान् कालेन युज्यति असत्यश्चाशुचिश्चैव हिंसा चैवाथ निर्घृणा असत्यादि चतुष्पादः सर्वांशः कामरूपधृक् नास्तिक्यलक्ष्मीर्दुःसङ्गो वेदबाह्यध्वनिः सदा क्रोधसङ्घकृष्णवर्णो महामहिषवेशवान् तावान्महेश्वरः प्रोक्तस्तिरोधास्तावदेव हि तदर्वाकर्मभोगो हि तदूर्ध्वं ज्ञानभोगकं तदर्वाकर्ममाया हि ज्ञानमाया तदूर्ध्वकं मा लक्ष्मीः कर्मभोगो वै याति मायेति कथ्यते मा लक्ष्मीर्ज्ञानभोगी वै याति मायेति कथ्यते तदूर्ध्वं नित्यभोगो हि तदर्वाङ्नश्वरं विदुः तदर्वाक्च तिरोधानं तदूर्ध्वं न हि बन्धनं तदर्वाक्पाशबन्धो हि तदूर्ध्वं न हि बन्धनं तदर्वाक्परिवर्तन्ते काम्यकर्मानुसारिणः निष्कामकर्मभोगस्तु तदूर्ध्वं परिकीर्तितः तदर्वाक्परिवर्तन्ते बिन्दुपूजापरायणाः तदूर्ध्वं हि व्रजन्त्येव निष्कामालिङ्गपूजकाः तदर्वाक्परिवर्तन्ते शिवान्यसुरपूजकाः शिवैकनिरता ये च तदूर्ध्वं सम्प्रयान्ति ते तदर्वाग्जीवकोटि स्यात् तदूर्ध्वं परकोटिका सांसारिका तदर्वाक्च मुक्ता खलु तदूर्ध्वकाः तदर्वाक्परिवर्तन्ते प्राकृतद्रव्यपूजकाः तदूर्ध्वं हि व्रजन्त्येते पौरुषद्रव्यपूजकाः तदर्वाक्शक्तिलिङ्गं तु शिवलिङ्गं तदूर्ध्वकम् तदर्वाग् आवृतं लिङ्गं तदूर्ध्वं हि निरावृतिं तदर्वाकल्पितं लिङ्गं तदूर्ध्वं वै न कल्पितं तदर्वाग् बाह्यलिङ्गं स्यात् अतरङ्गं तदूर्ध्वकं तदर्वाक्शक्तिलोका हि शतं वै द्वादशाधिकं तदर्वाग्बिन्दुरूपं हि नादरूपं तदुत्तरं तदर्वाकर्मलोकस्तु तदूर्ध्वं ज्ञानलोककः नमस्कारस्तदूर्ध्वं हि मदाहंकारनाशनः जनिजं वैति रोधानम् नानिषध्यायते इति ज्ञानशब्दात् एवं हि तिरोधाननिवारणात् तदर्वाक् परिवर्तन्ते ह्यादिभौतिकपूजकाः आध्यात्मिकार्चका एव तदूर्ध्वं सम्प्रयान्ति वै तावद्वै वेदिभागं तन् महालोकात्मलिङ्गके प्रकृत्या ज्येष्ठबन्धोऽपि वेद्यन्ते सम्प्रतिष्ठितः एवमेतादृशं ज्ञेयं सर्वं लौकिकवैदिकम् अधर्ममहिषारूढं कालचक्रं तरन्ति ते सत्यादिधर्मयुक्ता ये शिवपूजापराश्च ये तदूर्ध्वं वृषभो धर्मो ब्रह्मचर्यस्वरूपधृक् सत्यादिपादयुक्तस्तु शिवलोकाग्रदस्थितः क्षमाशृङ्गशमश्रोत्रो वेदध्वनिविभूषितः आस्तिक्यचक्षुर्निश्वास गुरुबुद्धिमना वृषः क्रियादिवृषभा ज्ञेयाः कारणादिषु सर्वदा तं क्रियावृषभं धर्मं कालातीतो अभितिष्ठति ब्रह्मविष्णुमहेशानां स्वस्वायुर्दिनमुच्यते तदूर्ध्वं न दिनं रात्रिर्न जन्म मरणादिकं पुनः कारणसत्यान्ता कारणब्रह्मणस्तथा गन्धाभिभ्यस्तु भूतेभ्यस्तदूर्ध्वं निर्मिताः सदा
सूक्ष्मगन्धस्वरूपाहि तिथा लोका चतुर्दश पुनः कारण विष्णोर्वै तिथा लोका चतुर्दश पुनः कारण रुद्रस्य लोकाष्टाविंशकामताः पुनश्च कारणेशस्य षट्पञ्चाशत्तदूर्धकाः ततः परं ब्रह्मचर्य लोकाख्यं शिवसम्मतम् तत्रैव ज्ञानकैलासे पञ्चावरण संयुते पञ्चमण्डल संयुक्तम् पञ्चब्रह्मकलान्वितम् आदिशक्ति समायुक्तम् आदिलिङ्गम् तु तत्र वै शिवालयमिदम् प्रोक्तम् शिवस्य परमात्मनः परशक्त्या समायुक्तस्तत्रैव परमेश्वरः सृष्टिस्थितिश्च संहारस्थिरो भावो अप्यनुग्रहः पञ्चकृत्य प्रवीणोऽसौ सच्चिदानन्द विग्रहः ध्यानधर्मः सदा यस्य सदानुग्रह तत्परः समाध्यासानम्यासीनः स्वात्मा रामो विराजते तस्य सन्दर्शनम् साध्यम् कर्मध्यानादिभिक्रमात् नित्यादिकर्मयजनात् शिवकर्म मतिर्भवेत् क्रियादिशिवकर्मभ्यः शिवज्ञानम् प्रसाधयेत् तद्दर्शनगताः सर्वे मुक्ता एव न संशयः मुक्तिरात्मस्वरूपेण स्वात्मा रामत्वमेव हि क्रियातपो जपज्ञान ध्यानधर्मेषु सुस्थितः शिवस्य दर्शनम् लब्ध्वा स्वात्मा रामत्वमेव हि यथा रविस्वकिरणाद् अशुद्धिम् अपनेष्यति कृता कृपा विचक्षणः शम्भुरज्ञानम् अपनेष्यति अज्ञानविनिवृत्तौ तु शिवज्ञानम् प्रवर्तत शिवज्ञानात् स्वस्वरूपम् आत्मा रामत्वमेष्यति आत्मा रामत्वसंसिद्धौ कृतकृत्यो भवे नरः पुनश्च शतलक्षेण ब्रह्मणः पदमाप्नुयात् पुनश्च शतलक्षेण विष्णोः पदमवाप्नुयात् पुनश्च शतलक्षेण रुद्रस्य पदमाप्नुयात् पुनश्च शतलक्षेण ऐश्वर्यम् पदमाप्नुयात् पुनश्चैवम् विधेनैव जपेन सुसमाहितः शिवलोकादिभूतम् हि कालचक्रमवाप्नुयात् कालचक्रम् पञ्चचक्रम् एकैकेन क्रमोत्तरे दृष्टिमोहौ ब्रह्मचक्रम् भोगमोहौ तु वैष्णवम् कोपमोहौ रौद्रचक्रम् भ्रमणम् चैश्वरम् विदुः शिवचक्रम् ज्ञानमोहौ पञ्चचक्रम् विदुर्बुधाः पुनश्च दशकोट्या हि कारणब्रह्मणः पदम् पुनश्च दशकोट्या हि तत्परदैश्वर्यमाप्नुयात् एवम् क्रमेण विश्वादेः पदम् लब्ध्वा महौजतः क्रमेण तत्पदैश्वर्यम् लब्ध्वा चैव महात्मनः शतकोटिमनुम् जप्त्वा पञ्चोत्तरमदन्द्रितः शिवलोकमवाप्नोति पञ्चम् आवरणाद्बहिः राजसम् मण्डपम् तत्र नदी संस्थानमुत्तमम् तपोरूप च वृषभस्तत्रैव परिदृश्यते सद्यो जातसि तत्स्थानम् पञ्चमावरणम् वरम् वामदेवसि च स्थानम् चतुर्थावरणम् पुनः अघोरनिलयम् पश्चात् तृतीयावरणम् परम् पुरुषस्यैव साम्बस्य द्वितीयावरणम् शुभम् ईशानस्य परस्यैव प्रथमावरणम् ददः ध्यानधर्मसि च स्थानम् पञ्चमम् मण्डपम् ददः बलिनाथस्य संस्थानम् तत्र पूर्णामृतप्रदम् चतुर्थम् मण्डपम् पश्चात् चन्द्रशेखरमूर्तिमत् सोमास्कन्दस्य च स्थानम् तृतीयम् मण्डपम् परम् द्वितीयम् मण्डपम् नृत्यमण्डपम् प्राहुरास्तिकाः प्रथमम् मूलमायायाः स्थानम् तत्रैव शोभनम् ततः परम् गर्भगृहम् लिङ्गस्थानम् परम् शुभम् नन्दिसंस्थानतः पश्चान्न विदुः शिववैभवम् नन्दीश्वरो बहिस्तिष्ठन् पञ्चाक्षरमुपासते एवम् गुरुक्रमाल्लब्धम् नन्दीशाच्च मया पुनः ततः परम् सुसंवेद्यम् शिवेनैवानुभावितम् शिवस्य कृपया साक्षात् शिवलोकस्य वैभवम् विज्ञातुम् शक्यते सर्वैर्नान्यथेत्याहुरास्तिकाः एवम् क्रमेण मुक्तास्युर्ब्राह्मणा वैजितेन्द्रियाः अन्येषाम् च क्रमम् वक्ष्ये गततः सुनुतादरात् गुरूपदेशाज्जाप्यम् वै ब्राह्मणानाम् नमोऽन्तिकम् पञ्चाक्षरम् पञ्चलक्षम् आयुष्यम् प्रजपेद्विधिः स्त्रीत्वापनयनार्थम् तु पञ्चलक्षम् जपेत् पुनः मन्त्रेण पुरुषो भूत्वा क्रमान्मुक्तो भवेद्बुधः क्षत्रियः पञ्चलक्षेण क्षत्रत्वम् अपनेष्यति पुनश्च पञ्चलक्षेण क्षत्रियो ब्राह्मणो भवेत् मन्त्रसिद्धिर्जपाचैव क्रमान्मुक्तो भवेन्नरः वैश्यस्तु पञ्चलक्षेण वैश्यत्वम् अपनेष्यति पुनश्च पञ्चलक्षेण मन्त्रक्षत्रिय उच्यते पुनश्च पञ्चलक्षेण क्षत्रत्वम् अपनेष्यति पुनश्च पञ्चलक्षेण मन्त्रब्राह्मण उच्यते शूद्रश्चैव नमोऽन्तेन पञ्चविंशतिलक्षदः मन्त्रविप्रत्वमापद्य पश्चात् शुद्धो भवेद्विजः नारी वाधनरो वाध ब्राह्मणो वान्य एव वा नमोऽन्तम् वा नमापूर्वम् आधुरः सर्वदा जपेत् तत्र स्त्रीणाम् तथैवोह्य गुरुर् निर्दर्शयेत्क्रमात् साधकः पञ्चलक्षान्ते
शिव प्रीत्यर्थमेव हि महाभिषेक नैवेद्यं कृत्वा भक्तां च पूजयेत्। पूजया शिव भक्तस्य शिव प्रीततरो भवेत्। शिवस्य शिव भक्तस्य भेदो नास्ति शिवो हि सः। शिव स्वरूपमन्त्रस्य धारणा शिव एव हि। शिव भक्त शरीरे हि शिवे तत्परमो भवेत्। शिव भक्ता क्रिया सर्व वेद सर्वक्रिया विदुः। यावद् तावत् शिवमन्त्रं येन जप्तं भवेत् क्रमात् तावद्वै शिवसान्निध्यं तस्मिन् देहेन संशयः। देवी लिङ्गं भवेद् रूपं शिवभक्तस्त्रियास्तथा। यावन्मन्त्रं जपे देव्यास्तावत् सान्निध्यमस्ति हि। शिवं सम्पूजये भीमान् स्वयं वै शब्दरूपभाक् स्वयं चैव शिवो भूत्वा परां शक्तिं प्रपूजयेत्। शक्तिं वेरं च लिङ्गं च ह्यालेख्या माययां यजेत्। शिवलिङ्गं शिवं मत्वा स्वात्मानं शक्तिरूपकं शक्तिलिङ्गं च देवीं च मत्वा स्वं शिवरूपकं शिवलिङ्गं नादरूपं बिन्दुरूपं च शक्तिकम् उपप्रधानभावेन अन्योन्यासक्तलिङ्गकं पूजये च शिवं शक्तिं स शिवो मूलभावनात्। शिवभक्तान् शिवमन्त्र रूपकान् शिवरूपकान् षोडशैरुपचारैश्च पूजयेद् इष्टमाप्नुयात्। येन शुश्रूषनादी च शिवभक्तस्य लिङ्गिनः आनन्दं जनयेद् विद्वान् शिवः प्रीततरो भवेत्। शिवभक्तान् स पत्नीकान् पत्न्या सह सदैव तत् पूजयेद् भोजनाद्यैश्च पञ्च वा दश वा शतं धने देहे च मन्त्रे च भावनायाम् अवञ्चकः। शिवशक्तिस्वरूपेण न पुनर्जायते भुवि। दाभेरथो ब्रह्मभागम् आकच्छं विष्णुभागकम् मुखं लिङ्गमिति प्रोक्तं शिवभक्तशरीरिकं मृतान् दाहादियुक्तान् वा दाहादिरहितान् मृतान् उद्दिश्य पूजयेद् आदिपितरं शिवमेव हि। पूजां कृत्वादिमातुश्च शिवभक्तांश्च पूजयेत्। पितृलोकं समासाद्य क्रमान्मुक्तो भवेन्मृतः। क्रियायुक्तदशभ्यश्च तपोयुक्तो विधिष्यते। तपोयुक्तशतेभ्यश्च जपयुक्तो विधिष्यते। जपयुक्तसहस्रेभ्यः शिवज्ञानी विधिष्यते। शिवज्ञानिषु लक्षेषु ध्यानयुक्तो विधिष्यते। ध्यानयुक्तेषु कोटिभ्यः समाधिस्थो विधिष्यते। उत्तरोत्तरवैशिष्ट्यात् पूजायामुत्तरोत्तरं फलं वैशिष्ट्यरूपं च फलं वैशिष्ट्यरूपं च दुर्विज्ञेयं मनीषिभिः। तस्माद्वै शिवभक्तस्य माहात्म्यं वेति को नरः। शिवशक्त्यो पूजनं च शिवभक्तस्य पूजनं कुरुते यो नरो भक्त्या स शिवः शिव मेधते। य इमं भटतेऽध्यायम् अथर्वद्वेदसम्मतं शिवज्ञानी भवेदिप्रह शिवेन सह मोदते। श्रावये शिवभक्तांश्च विशेषज्ञो मुनीश्वराः। शिवप्रसादसिद्धिः स्यात् शिवस्य कृपया बुधाः। इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां सप्तदशोऽध्यायः। ओम् इति वरलियो विद्येश्वरसंहितैल 17வது அத்தியாயம் பூர்த்தி பண்ணியிருக்கு. அடுத்து 18வது அத்தியாயம். ஓம். ஓம் ஸ்ரீ சிவமகாபுராணத்துடைய தொடர்ச்சி வித்யேஸ்வர சம்ஹிதா 18வது அத்தியாயம் இப்போ ஆரம்பம். ஓம் அத அஷ்டாதசோத்யாயஹ बन्धमोक्षस्वरूपं शिवलिङ्गमाहात्म्यं च ऋषयवूचुः। बन्धमोक्षस्वरूपं हि ब्रूहि सर्वार्थवित्तम। सूत उवाच बन्धं मोक्षं तथोपायं वक्ष्येऽहं शृणुतादरात्। प्रकृत्याद्यष्टबन्धेन बद्धो जीवस्स उच्यते। प्रकृत्याद्यष्टबन्धेन निर्मुक्तो मुक्त उच्यते। प्रकृत्यादिवशीकारो मोक्ष इत्युच्यते स्वतः। बद्धजीवस्तु निर्मुक्तो मुक्तजीवस्य कथ्यते। प्रकृत्यग्रे ततो बुद्धिरहंकारो गुणात्मकः। पञ्चतन्मात्रमित्येतत् प्रकृत्याद्यष्टकं विदुः। प्रकृत्याद्यष्टजो देहो देहजं कर्म उच्यते। पुनश्च कर्मजो देहो जन्म कर्म पुनः पुनः। शरीरं त्रिविधं ज्ञेयं स्थूलं सूक्ष्मं च कारणं। स्थूलं व्यापारदं प्रोक्तं सूक्ष्मम् इन्द्रियभोगदं। कारणं त्वात्मभोगार्थं जीवकर्मानुरूपदः। सुखं दुःखं पुण्यपापैः कर्मभिः फलमश्नुते। तस्माभिकर्मरज्ज्वाहि बद्धो जीवः पुनः पुनः। शरीरत्रयकर्मभ्यां चक्रवद्भ्राम्यते सदा। चक्रभ्रमणनिवृत्त्यर्थं चक्रकर्तारमीडयेत्। प्रकृत्यादिमहाचक्रं प्रकृतेः परतः शिवः।
चक्रकर्ता महेशो हि प्रकृते परतो यदह पिबति बाध वदमति जीवन बालो जलम यथा शिवस्तथा प्रकृत्यादि वशीकृत्याधितिष्ठति सर्वं वशीकृतं यस्मात् तस्मात् शिव इति स्मृतः शिव एव हि सर्वज्ञः परिपूर्णश्च निःस्पृहः सर्वज्ञता तृप्तिरनादिबोधः स्वतंत्रता नित्यमलुप्तशक्तिः अनन्तशक्तिश्च महेश्वरस्य यन्मानसैश्वर्यमवैति वेदः अतः शिवप्रसादेन प्रकृत्यादिवशं भवेद् शिवप्रसादलाभार्थं शिवमेव प्रपूजयेद् निःस्पृहस्य च पूर्णस्य तस्य पूजा कथं भवेद् शिवोद्देशकृतं कर्म प्रसादजनकं भवेद् लिङ्गेधेरे भक्तजने शिवमुद्दिश्य पूजयेद् कायेन मनसा वाचा धनेनापि प्रपूजयेद् पूजयादु महेशो हि प्रकृतः परमः शिवः प्रसादं कुरुते सत्यं भोजकस्य विशेषतः शिवप्रसादात् कर्माद्यं क्रमेण स्ववशं भवेद् कर्मारभ्य प्रकृत्यन्तं यदा सर्वं वशं भवेद् तदा मुक्त इति प्रोक्त स्वात्मा रामो विराजते प्रसादात् परमेशस्य कर्म देहो यदा वशः तदा वै शिवलोके तु वासः सालोक्यमुच्यते सामीप्यं यान्ति साम्बस्य तन्मात्रे च वशं गते तदा तु शिवसायुज्यम् आयुधाद्यैः क्रियादिभिः महाप्रसादलाभे च बुद्धिश्चापि वशा भवेत् बुद्धिस्तु कार्यं प्रकृते तत्सार्ष्टिर् इति कथ्यते पुनर्महाप्रसादेन प्रकृतिर्वशमेष्यति शिवस्य मानसैश्वर्यं तदा यत्नं भविष्यति सार्वज्ञाद्यं शिवैश्वर्यं लब्ध्वा स्वात्मनि राजते तत्सायुज्यमिति प्राहुर्वेदागमपरायणाः एवं क्रमेण मुक्तिस्याद् लिङ्गादौ पूजया स्वतः अतः शिवप्रसादार्थं क्रियाद्यैः पूजयेत् शिवं शिवक्रिया शिवतपः शिवमन्त्रजपः सदा शिवज्ञानं शिवध्यानम् उत्तरोत्तरमभ्यसेत् आसुते रामृते कालं नयेद्वै शिवचिन्तया सद्यादिभिश्च कुसुमैरर्चयेत् शिवमेष्यति ऋषयवूचुः लिङ्गादौ शिवपूजाया विधानं ब्रूहि सुव्रत सूत उवाच लिङ्गानां च क्रमं वक्ष्ये यथावत् शृणुतद्विजाः तदेव लिङ्गं प्रथमं प्रणवं सार्वकामिकम् सूक्ष्मप्रणवरूपं हि सूक्ष्मरूपं तु निष्कलं स्थूललिङ्गं हि सकलं तत्पञ्चाक्षरमुच्यते तयोः पूजा तपः प्रोक्तं साक्षान् मोक्षप्रदे उभे पौरुषप्रकृतिभूतानि लिङ्गानि सुबहूनि च तानि विस्तरतो वक्तुं शिवो वेत्ति न चापरः भूविकारानि लिङ्गानि ज्ञातानि प्रब्रवीमिवः स्वयंभुलिङ्गं प्रथमं बिन्दुलिङ्गं द्वितीयकं प्रतिष्ठितं चरं चैव गुरुलिङ्गं तु पञ्चमम् देवर्षितपसा तुष्टः सान्निध्यार्थं तु तत्र वै पृथिव्यन्तर्गतः शर्वो बीजं वै नादरूपदः स्थावराङ्गुरवद्भूमिम् उद्भिद्य व्यक्तयेवदः स्वयंभूतं जातमिति स्वयंभूरिति तं विदुः तल्लिङ्गपूजया ज्ञानं स्वयमेव प्रवर्धते सुवर्णरजतादौ वा पृथिव्यां स्तण्डिरेऽपि वा स्वहस्ताल्लिखितं लिङ्गं शुद्धप्रणवमन्त्रकम् यन्त्रलिङ्गं समालिख्य प्रतिष्ठावाहनं चरेत् बिन्दुनादमयं लिङ्गं स्थावरं जङ्गमं जयत् भावनामयमेतद्धि शिवदृष्टं न संशयः यत्र विश्वस्य देशम्भुस्तत्र तस्मै फलप्रदः स्वहस्ताल्लिखिते यन्त्रे स्थावरात् आवकृत्रिमे आवाह्य पूजयेच्छम्भं षोडशैर् उपचारकैः त्वमैश्वर्यमाप्नोति ज्ञानमभ्यासतो भवेत् देवैजर्षिभिश्चापि स्वात्मसिद्ध्यर्थमेव हि समन्त्रेणात्महस्तेन कृतं यच्छुद्धमण्डले शुद्धभावनया चैव स्थापितं लिङ्गमुत्तमं तल्लिङ्गं पौरुषं प्राहुस्तत्प्रतिष्ठितमुच्यते तल्लिङ्गं पूजया नित्यं पौरुषैश्वर्यमाप्नुयात् महद्भिर्ब्राह्मणैश्चापि राजभिश्च महाधनैः शिल्पिना कल्पितं लिङ्गं मन्त्रेण स्थापितं जयत् प्रतिष्ठितं प्राकृतं हि प्राकृतैश्वर्यभोगदम् यदूर्जितं च नित्यं च तद्धि पौरुषमुच्यते यद्दुर्बलमनित्यं च तद्धि प्राकृतमुच्यते लिङ्गं नाभिस्तदा जिह्वा नासाग्रं च शिखाक्रमात् कट्यादिषु त्रिलोकेषु लिङ्गमाध्यात्मिकं चरं पर्वतं पौरुषं प्रोक्तं भूतलं प्राकृतं विदुः वृक्षादिपौरुषं ज्ञेयं गुल्मादि प्राकृतं विदुः पाष्टिकं प्राकृतं ज्ञेयं शालीगोधूमपौरुषम् ऐश्वर्यं पौरुषं विद्यात् अणिमाद्यष्टसिद्धिदम् सुस्त्रीधनादिविषयं प्राकृतं प्राहुरास्तिकाः प्रथमं चरलिङ्गेषु रसलिङ्गं प्रकथ्यते रसलिङ्गं ब्राह्मणानां सर्वाभीष्टप्रदं भवेत् बाणलिङ्गं क्षत्रियाणां महाराज्यप्रदं शुभं स्वर्णलिङ्गं तु वैश्यानां महाधनपतिस्त्वदं शिलालिङ्गं तु शूद्राणां महाशुद्धिकरं शुभं
स्फाटिकं बाणलिङ्गं च सर्वेषां सर्वकामदं स्वीयाभावेन्यदीयं तु पूजायां न निषिध्यते। श्रीनां तु पार्थिवं लिङ्गं स भर्तॄणां विशेषतः विधवानां प्रवृत्तानां स्फाटिकं परिकीर्तितं विधवानां प्रवृत्तानां रथलिङ्गं विधिष्यते। बाल्ये वा यौवने वापि वार्धके वापि सुव्रताः शुद्धस्फटिकलिङ्गं तु स्त्रीणां सत्सर्वभोगदं प्रवृत्तानां पीठपूजा सर्वाभीष्टप्रदा भुवि। पात्रेणैव प्रवृत्तस्तु सर्वपूजा समाचरेत्। अभिषेकान्ते च नैवेद्यं शाल्यन्नेन समाचरेत्। पूजान्ते स्थापये लिङ्गं सम्पुटेषु पृथग्गृहे। करपूजा निवृत्तानां सुभोज्यं तु निवेदयेत्। निवृत्तानां परं सूक्ष्मं लिङ्गं मेव विधिष्यते। विभूत्यभ्यर्चनं कुर्या विभूतिं च निवेदयेत्। पूजां कृत्वा ततल्लिङ्गं शिरसा धारयेत् सदा। विभूतित्रिविधा प्रोक्ता लोकवेदशिवाग्निभिः। लोकाग्निजमधोभस्म द्रव्यशुद्ध्यर्थम् आवहेत्। मृद्दारुलोहरूपाणां धान्यानां च तथैव च तिलादीनां च द्रव्याणां वस्त्रादीनां तथैव च तथा पर्युषितानां च भस्मना शुद्धिरिष्यते। श्वादिभिर्दूषितानां च भस्मना शुद्धिरिष्यते। सजलं निर्जलं भस्म यथा योग्यं तु योजयेत्। वेदाग्निजं तथा भस्म तत्कर्मान्तेषु धारयेत्। मन्त्रेण क्रियया जन्यं कर्माग्नो भस्मरूपधृक् तद्भस्मधारणात् कर्म स्वात्मन्यारोपितं भवेत्। अघोरेणात्ममन्त्रेण बिल्वकाष्ठं प्रदाहयेत्। शिवाग्निर् इति सम्प्रोक्तस्तेन दग्धं शिवाग्निजं कपिला गोमयं पूर्वं केवलं गव्यमेव वा शम्यश्वत्थपलाशान् वा वटारग्वद बिल्वकान् शिवाग्निना दहेच्छुद्धं तद्वै भस्म शिवाग्निजं। दर्भाग्नौ वा दहेत्काष्ठं शिवमन्त्रं समुच्चरन् सम्यक् संशोध्य वस्त्रेण नवकुम्भे निधापयेत्। दीप्त्यर्थं तत्तु सङ्ग्राह्यं मान्यते पूज्यतेऽपि च। भस्मशब्दार्थ एवं हि शिवः पूर्वं तथा करोत्। यथा स्वविषये राजा सारं गृह्णाति यत्करम् यथा मनुष्या सत्यादीन् दग्ध्वा सारं भजन्ति वै यथा हि जाठराग्निश्च भक्ष्यादीन् विविधान् बहून् दग्ध्वा सारतरं सारा स्वदेहं परिपुष्यति तथा प्रपञ्चकर्तापि स शिवः परमेश्वरः। स्वाधिष्ठेयप्रपञ्चस्य दग्ध्वा सारं गृहीतवान् दग्ध्वा प्रपञ्चं दग्धस्म स्वात्मन्यारोपयच्छिवः। उद्धूलनस्य व्याजेन जगत्सारं गृहीतवान् स्वरत्नं स्थापयामास स्वकीये हि शरीरके केशमाकाशसारेण वायुसारेण वै मुखम् हृदयं चाग्निसारेण त्वपां सारेण वै कटिं जानू चावनिसारेण तद्वत्सर्वं तदङ्गकं ब्रह्मविष्णोश्च रुद्राणां सार चैव त्रिपुण्ड्रकं तथा तिलकरूपेण ललाटान्ते महेश्वरः। भवृद्ध्या सर्वमेतद्धि मन्यते स्वयमित्यसौ प्रपञ्चसार सर्वस्वम् अनेनैव वशीकृतम् तस्मादस्य वशीकर्ता नास्तीति स शिवस्मृतः। यथा सर्वमृगाणां च हिंसको मृगसिंसहिंसकः अस्य हिंसामृगो नादि तस्मा सिंह इतीरितः। शं नित्यं सुखमानन्दम् इकारः पुरुषस्मृतः। वकारः शक्तिरमृतं मेलनं शिव उच्यते। तस्मादेवं स्वमात्मानं शिवं कृत्वार्चयेत् शिवं। तस्मादुद्धूलनं पूर्वं त्रिपुण्ड्रं धारयेत् परम्। पूजाकाले हि सजलं शुद्ध्यर्थं निर्जलं भवेत्। दिवा वा यदि वा रात्रौ नारी वा धनरोऽपि वा पूजातं सजलं भस्म त्रिपुण्ड्रेणैव धारयेत्। त्रिपुण्ड्रं सजलं भस्म धृत्वा पूजां करोति यः। शिवपूजाफलं साङ्गं तस्यैः सुनिश्चितं। भस्म वै शिवमन्त्रेण धृत्वा यत्याश्रमी भवेत्। शिवाश्रमीति सम्प्रोक्तः शिवैक परमो यदः। शिवव्रतैकनिष्ठस्य नाशौचं न च सूतकम् ललाटेऽग्नेऽसितं भस्मतिलकं धारयेन्मृदा। स्वहस्तात् गुरुहस्ताद्वा शिवभक्तस्य लक्षणं गुणान् रुन्ध इति प्रोक्तो गुरुशब्दस्य विग्रहं सविकारान् राजसादीन् गुणान् रुन्धेर्यपोहति। गुणातीतः परशिवो गुरुरूपं समाश्रितः गुणत्रयं व्यपोहाग्रे शिवं बोधयतीरितः। विश्वस्तानां तु शिष्यानां गुरुरित्यभिधीयते। तस्माद् गुरुशरीरं तु गुरुलिङ्गं भवेद्बुधः। गुरुलिङ्गस्य पूजा तु गुरुशुश्रूषणं भवेत्। हृदं करोति शुश्रूषा कायेन मनसा गिरा। उक्तं यद्गुरुणा पूर्वं शक्यं वा शक्यमेव वा करोत्येव हि पूतात्मा प्राणैरपि धनैरपि। तस्माद् वै शासने योग्यः शिष्य इत्यभिधीयते। शरीराद्यर्थकं सर्वं गुरो गत्वा सुशिष्यकः अग्रपाकं निवेद्याग्रे भुञ्जीयाद्गुर्वनुज्ञया।
शिष्यपुत्र इति प्रोक्त सदा शिष्यत्वयोगदः जिह्वालिंगान् मंत्रशुक्रं कर्णयोनो निशिच्य वै जातःपुत्रो मंत्रपुत्रः पितरं पूजयेद् गुरुं निमज्जयति पुत्रं वै संसारे जनकः पिता संतारयति संसारा गुरुर्वै बोधकः पिता उभयोरन्तरं ज्ञात्वा पितरं गुरुमर्चयेत् शृङ्गशुश्रूषया चापि धनादि स्वाजितैर्गुरुं पादादिकेश पर्यन्तं लिङ्गान्यङ्गानि यद्गुरोः धनरूपैः पादकादैः पादसङ्ग्रहनादिभिः स्नानाभिषेक नैवेद्यैर्भोजनैश्च प्रपूजयेत् गुरुपूजैव पूजा स्यात् शिवस्य परमात्मनः गुरुशेषं तु यत्सर्वम् आत्मशुद्धिकरं भवेत् गुरोशेष शिवोच्चिष्टं जलमन्नादिनिर्मितं शिष्यानां शिवभक्तानां ग्राह्यं भोज्यं भवेद्विजाः गुर्वनुज्ञाविरहितं चोरवाक् चोरवत्सकलं भवेत् गुरोरपि विशेषज्ञं यत्नान् गृह्णीत वै गुरुम् अज्ञानमोचनं साध्यं विशेषज्ञो हि मोचकः आदौ च विघ्नशमनं कर्तव्यं कर्म पूर्तये निर्विघ्नेन कृतं साङ्गं कर्म वै सफलं भवेत् तस्मात् सकलकर्मादौ विघ्नेशं पूजयेद्बुधः सर्वबाधानिवृत्त्यर्थं सर्वान् देवान् यजेद्बुधः ज्वरादि ग्रन्थिरोगा च बाधा ह्याध्यात्मिकी मता पिशाच जम्बुकादीनां वल्मीकाद्युद्भवे तथा अकस्मादेव गोधादिजन्तूनां पतनेऽपि च गृहे कच्छपसर्पस्त्री दुर्जनादर्शनेऽपि च वृक्षनारीकवादीनां प्रसूतिविषयेऽपि च भावी दुःखं समायाति तस्मात् ते भौतिका मताः अमेभ्या च निपातश्च महामारी तथैव च ज्वरमारीविसूचिश्च गोमारी च मसूरिका जन्मक्षग्रहसङ्क्रान्तिग्रहयोगाः स्वराशिके दुःस्वप्नदर्शनाद्या च मता वै ह्याभिरैविकाः शवचाण्डालपतितस्पर्शात् अन्तर्गृहे गते एतादृशे समुत्पन्ने भावि दुःखस्य सूचके शान्तियज्ञं तु मतिमान् कुर्यात् तद्दोषशान्तये देवालये ध गोष्ठे वा चैत्ये वापि गृहाङ्गने प्रदेशोन्नतं धिष्ण्ये वै द्विहस्ते च स्वलं कृते भारमात्रं व्रीहिधान्यं प्रस्थाप्य परिसृत्य च मध्ये विलिख्य कमलं तथा दिक्षु विलिख्य वै तन्तुना वेष्टितं कुम्भं नवगुग्गुलधूपितं मध्ये स्थाप्य महाकुम्भं तथा दिक्ष्वपि विन्यसेत् सनालाम्रककूर्चादीन् कलशां च तथाष्टसु पूरयेन्मन्त्रपूतेन पञ्चद्रव्यसुतेन हि प्रक्षिपेन्नवरत्नानि नीलादीन् क्रमशस्तथा कर्मजं कर्मज्ञं च सपत्नीकम् आचार्यं वरयेद्बुधः सुवर्णप्रतिमां विष्णोरिन्द्रादीनां च निक्षिपेत् तशिरस्के मध्यकुम्भे विष्णुमावाह्य पूजयेत् प्रागादिषु यथा मन्त्रम् इन्द्रादीन् क्रमशो यजेत् तत्तन्नाम्ना चतुर्थ्यां च नमोऽन्तेन यथाक्रमम् आवाहनादिकं सर्वम् आचार्येनैव कारयेत् आचार्यमृद्विजा सार्धं तन्मन्त्रान् प्रजपेच्छदम् कुम्भस्य पश्चिमे भागे जपान्ते होममाचरेत् कोटिं लक्षं सहस्रं वा शतमष्टोत्तरं बुधाः एकाहं वा नवाहं वा तथा मण्डलमेव वा यथा योग्यं प्रकुर्वीत कालदेशानुसारतः शमी होमश्च शान्त्यर्थे वृत्त्यर्थे च फलाशकं समिदन्नाज्यकैर्द्रव्यैर्नाम्ना मन्त्रेण बाहुनेत् प्रारम्भे यत्कृतं द्रव्यं तत्क्रियान्तं सर्वाचरेत् पुण्याहं वाचयित्वा ते दिने सम्प्रोक्षये जलैः ब्राह्मणान् भोजयेत्तश्चाद्यावदाहुतिसङ्ख्यया आचार्य च हविष्याशी ऋद्विजश्च भवेद्बुधाः आदित्यादीन् ग्रहानिष्ट्वा सर्वहोमान्त एव हि ऋद्विग्भ्यो दक्षिणां दद्यान् नवरत्नं यथा क्रमं दशदानं ददः कुर्याद् भूरिदानं ततः परं बालानाम् उपवीतानां गृहिणां वनिनां धनं कन्यानां च सभर्तॄणां विधवानां ततः परं तन्त्रोपकरणं सर्वम् आचार्याय निवेदयेत् उत्पादानां च मारीणां दुःखस्वामीयमस्मृतः तस्माद्यमस्य प्रीत्यर्थं कालदानं प्रदापयेत् शतनिष्केन वा कुर्याद् दशनिष्केन वा पुनः पाशां कृतधरं कालं कुर्याद् पुरुषरूपिणं तत्स्वर्णप्रतिमादानं कुर्याद् दक्षिणया सह तिलदानं दधः कुर्यात् पूर्णायुष्यप्रसिद्धये आज्यावेक्षणदानं च कुर्याद्व्याधिनिवृत्तये सहस्रं भोजयेद्विप्रां दरिद्रः शतमेव वा वित्ताभावे दरिद्रस्तु यथाशक्ति समाचरेत् भैरवस्य महापूजां कुर्यात् भूतादिशान्तये महाभिषेकं नैवेद्यं शिवस्यान्ते तु कारयेत् ब्राह्मणान् भोजयेत् पश्चात् भूरिभोजनरूपतः एवं कृतेन यज्ञेन दोषशान्तिमवाप्नुयात्
शांति यज्ञमिमं कुर्याद् वर्षे वर्षे तु फाल्गुणे दुर्दर्शनादौ सद्यो वै मास मात्रे समाचरेत् महापापादि संप्राप्तौ कुर्याद् भैरव पूजनम् महाव्याधिसमुत्पत्तौ संकल्पं पुनराचरेत् सर्वाभावे दरिद्रस्तु दीपदानमधाचरेत् तदप्यशक्तः स्नात्वा वै यत्किञ्चित् दानमाचरेत् दिवाकरं नमस्कुर्यात् मन्त्रे मन्त्रेण अष्टोत्तरं शतम् सहस्रमयुतं लक्षं कोटिं वा कारयेद्बुधः नमस्कारात्मयज्ञेन तुष्टास्युः सर्वदेवताः त्वत्स्वरूपेऽर्पिता बुद्धिर्न ते शून्ये च रोचते याचास्म्यद् अहं तेति त्वयि दृष्टे विवर्जिता नम्नोऽहं हि स्वदेहेन भो महां स्वमधिप्रभो न शून्यो मत्स्वरूपो वै तदधासोऽस्मि साम्प्रतम् यथा योग्यं स्वात्मयज्ञं नमस्कारं प्रकल्पयेत् अधात्र शिव नैवेद्यं दत्त्वा ताम्बूलमाहरेत् शिवप्रदक्षिणं कुर्यात् स्वयमष्टोत्तरं शतं सहस्रमयुतं लक्षं कोटिं मन्येन कारयेत् शिवप्रदक्षिणा सर्वं पादकं नश्यति क्षणात् दुःखस्य मूलं व्याधिर्हि व्याधेर्मूलं हि पादकं धर्मेनैव हि पापानाम् अपनोधनमीरितं शिवो देशकृतो धर्मः क्षमः पापविनोदने अध्यक्षं शिवधर्मेषु प्रदक्षिणमिदीरितं क्रियया जपरूपं हि प्रणवं तु प्रदक्षिणं जननं मरणं द्वन्द्वं मायाचक्रमिदीरितं शिवस्य मायाचक्रे हि बलिपीठं तदुच्यते बलिपीठं समारभ्य प्रादक्षिण्यक्रमेण वै पदे पदान्तरं गत्वा बलिपीठं समाविशेत् नमस्कारं ददकुर्या प्रदक्षिणमिदीरितं निर्गमा जननं प्राप्तं नमस्त्वात्मसमर्पणं जननं मरणं द्वन्द्वं शिवमाया समर्पितं शिवमायार्पितद्वन्द्वो न पुनस्त्वात्मभाग्भवेत् यावद्देहं क्रियाधीन सजीवो बद्ध उच्यते देहत्रयवशीकारे मोक्ष इत्युच्यते बुधैः मायाचक्रप्रणेता हि शिवः परमकारणं शिवमायार्पितद्वन्द्वं शिवस्तु परिमार्जति शिवेन कल्पितं द्वन्द्वं तस्मिन्नेव समर्पयेत् शिवस्यादिप्रियं विद्या प्रदक्षिणं नमो बुधाः प्रदक्षिणनमस्काराः शिवस्य परमात्मनः षोडशैरुपचारैश्च कृता पूजा फलप्रदा प्रदक्षिणानि विनाश्यं हि पादकं नास्ति भूतले प्रदक्षिणाविनाश्यं हि पादकं नास्ति भूतले तस्मात् प्रदक्षिणेनैव सर्वपापं विनाशयेत् शिवपूजा परो मौनी तस्य सत्यादिगुणसंयुतः क्रियातपोजपज्ञान ध्यानेष्वैकैकमाचरेत् ऐश्वर्यं दिव्यदेहश्च ज्ञानम् अज्ञानसंशयः शिवसान्निध्यमित्येतत् क्रियादीनां फलं भवेत् करणेन फलं यादि तमसः परिहापनात् जन्मनः परिमार्जित्वाद्यमुद्ध्या जनितानिव यथा देशं यथा कालं यथा देहं यथा धनं यथा योग्यं प्रकुर्वीत क्रियादीं शिवभक्तिमान् न्यायाजितं सुवित्तेन वधेत् प्राज्ञशिवस्थले जीवहिंसादिरहितम् अतिक्लेशविवर्जितम् पञ्चाक्षरेण जप्तं च तोयमन्नं विदुःसुखम् अथवाहुर्दरिद्रस्य भिक्षान्नं ज्ञानदं भवेद् शिवभक्तस्य भिक्षान्नं शिवभक्तिविवर्धनम् शम्भुसत्रमिति प्राहुर्भिक्षान्नं शिवयोगिनः येन केनापि उपायेन यत्र कुत्रापि भूतले शुद्धा न भुक्सदा मौनी रहस्यं न प्रकाशयेत् प्रकाशयेत्तु भक्तानां शिवमाहात्म्यमेव हि रहस्यम् शिवमन्त्रस्य शिवो जानाति नापरः शिवभक्तो वसेन्नित्यं शिवलिङ्गं समाश्रितः स्थाणुलिङ्गाश्रयेणैव स्थाणुर्भवति भूसुराः पूजयाचरलिङ्गस्य क्रमान्मुक्तो भवे ध्रुवम् सर्वमुक्तं समासेन साध्यसाधनमुत्तमम् व्यासेन यत्पुरा प्रोक्तम् यच्छ्रुतं हि मया पुरा भद्रम् अस्तु हिवोऽस्माकम् शिवभक्तिर्दृढास्तु सा य इमं भटतेऽध्यायम् यः शृणोति नरः सदा शिवज्ञानं स लभते शिवस्य कृपया बुधाः इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां साध्यसाधनखण्डे शिवलिङ्गमाहात्म्यवर्णनं नाम अष्टादशोऽध्यायः ओम् ओम् अथ एकोनविंशोऽध्यायः पार्थिवपूजनमाहात्म्यं भस्मप्रकाराभिधानं च ऋषयवूचुः सूतसूतचिरं जीवधन्यस्त्वं शिवभक्तिमान् सम्यगुक्तस्त्वया लिङ्गमहिमा सत्फलप्रदः यत्र पार्थिवमाहे च लिङ्गस्य महिमाधुना सर्वोत्कृष्टश्च कथितो व्यासतो ब्रूहितं पुनः सूत उवाच शृणुध्वं ऋषयः सर्वे सद्भक्त्या आदरतोऽखिलाः शिवपार्थिवलिङ्गस्य महिमा प्रोच्यते मया उक्ते श्वेतेषु लिङ्गेषु
पार्थिवं लिंगमुत्तमं तस्य पूजनतो विप्रा बहवः सिद्धिमागताः हरिर्ब्रह्माज ऋषयः तत्प्रजापतयस्तथा सम्पूज्य पार्थिवं लिंगं प्रापुः सर्वे प्सितं द्विजाः देवासुरमनुष्याश्च गन्धर्वोरगराक्षसाः अन्येऽपि बहवस्तं सम्पूज्य सिद्धिं गताः पराम् कृते रत्नमयं लिंगं त्रेतायां हेमसंभवं द्वापरे पारदं श्रेष्ठं पार्थिवं तु कलवयुगे अष्टमूर्तिषु सर्वासु मूर्तिर्वै पार्थिवी वरा अनन्यपूजिता विप्रा ततस्तस्मान् महत्फलं यथा सर्वेषु देवेषु ज्येष्ठः श्रेष्ठो महेश्वरः एवं सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते यथा नदीषु सर्वासु ज्येष्ठा श्रेष्ठासुरापगा तथा सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते यथा सर्वेषु मन्त्रेषु प्रणवो हि महान् स्मृतः तथेदं पार्थिवं श्रेष्ठम् आराध्यं पूज्यमेव हि यथा सर्वेषु वर्णेषु ब्राह्मणः श्रेष्ठ उच्यते तथा सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते यथा पुरीषु सर्वासु काशी श्रेष्ठतमा स्मृता तथा सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते यथा व्रतेषु सर्वेषु शिवरात्रिव्रतं परं तथा सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते यथा देवीषु सर्वासु शैवी शक्तिः परा स्मृता तथा सर्वेषु लिंगेषु पार्थिवं श्रेष्ठमुच्यते प्रकृत्य पार्थिवं लिंगं योऽन्यदैवं प्रपूजयेत् वृथा भवति सा पूजा स्नानदानादिकं वृथा पार्थिवाराधनं पुण्यं धन्यम् आयुविवर्धनम् तुष्टिदं पुष्टिदं श्रीदं कार्यं साधकसत्तमैः यथा लब्धोपचारी च भक्तिश्रद्धा समन्वितः पूजयेत् पार्थिवं लिंगं सर्वकामार्थसिद्धिदं यः कृत्वा पार्थिवं लिंगं पूजयेत् शुभवेदिकम् इहैव धनवान् श्रीमानन्दे रुद्रो अभिजायते त्रिसन्ध्यं योऽर्चयेल्लिङ्गं कृत्वा बिल्वेन पार्थिवं दशैकादशकं यावत् तस्य पुण्यफलं शृणु अनेनैव स्वदेहेन रुद्रलोके महीयते पापहं सर्वमर्त्यानां दर्शनास्पर्शनादपि जीवन्मुक्तः स वै ज्ञानी शिव एव न संशयः तस्य दर्शनमात्रेण भुक्तिर्मुक्तिश्च जायते शिवं ह्यः पूजयेन्नित्यं कृत्वा लिङ्गं तु पार्थिवम् यावज्जीवनपर्यन्तं सयाति शिवमन्दिरं मृडेनाम् अप्रमितान् वर्षान् शिवलोके हि तिष्ठति सकामः पुनरागत्य राजेन्द्रो भारते भवेत् निष्कामः पूजयेन्नित्यं पार्थिवं लिङ्गमुत्तमम् शिवलोके सदा तिष्ठे तस्य सायुज्यमाप्नुयात् पार्थिवं शिवलिङ्गं च विप्रो यदि न पूजयेत् सयादि नरकं घोरं शूलप्रोतं सुदारुणं यथा कथंचिद्विधिना रम्यं लिङ्गं प्रकारयेत् पञ्चसत्र विधानं च पार्थिवेन विचारयेत् अखण्डं दद्धि कर्तव्यं न विखण्डं प्रकारयेत् विखण्डं तु प्रकुर्वाणो नैव पूजाफलं लभेत् रत्नजं हेमजं लिङ्गं पारदं स्फाटिकं तथा पार्थिवं पुष्परागोत्तम् अखण्डं तु प्रकारयेत् अखण्डं तु चरं लिङ्गं द्विखण्डम् अचरं स्मृतं खण्डाखण्डविचारोऽयं सचराचरयो स्मृतः वेदिका तु महाविद्या लिङ्गं देवो महेश्वरः अतो हि स्थावरे लिङ्गे स्मृता श्रेष्ठा द्विखण्डता द्विखण्डं स्थावरं लिङ्गं कर्तव्यं हि विधानतः अखण्डं जङ्गमं प्रोक्तं शैव सिद्धान्तवेदिभिः द्विखण्डं तु चरं लिङ्गं कुर्वन्त्यज्ञानमोहिताः नैव सिद्धान्तवेत्तारो मुनयः शास्त्रकोविदाः अखण्डं स्थावरं लिङ्गं द्विखण्डं चरमेव च ये कुर्वन्ति नरा मूढा न पूजा फलभागिनः तस्माच्छास्त्रोक्तविधिना अखण्डं चरसंज्ञकं द्विखण्डं स्थावरं लिङ्गं कर्तव्यं परया मुदा अखण्डे तु चरे पूजा सम्पूर्णफलदायिनी द्विखण्डे तु चरे पूजा महाहानिप्रदा स्मृता अखण्डे स्थावरे पूजा न कामफलदायिनी प्रत्यवायकरी नित्यं इत्युक्तं शास्त्रवेदिभिः इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां साध्यसाधनखण्डे पार्थिवशिवलिङ्गपूजनमाहात्यवर्णनं नाम एकोनविंशोऽध्यायः ॐ अथ विंशोऽध्यायः वैदिकः पार्थिवपूजनप्रकारः सूत उवाच अथ वैदिकभक्तानां पार्थिवार्चा निगद्यत वैदिकेनैव मार्गेण भुक्तिमुक्तिप्रदायिनी सूत्रोक्तविधिना स्नात्वा सन्ध्यां कृत्वा यथाविधि ब्रह्मयज्ञं विधायादौ ततस्तर्पणमाचरेत् नैतिकीं सकलं कामं विधायानन्तरं पुमान् शिवस्मरणपूर्वं हि भस्मरुद्राक्षधारकः वेदोक्तविधिना सम्यक् सम्पूर्णफलसिद्धये पूजयेत् परया भक्त्या पार्थिवं लिङ्गमुत्तमं नदीतीरे तडागे च पर्वते काननेऽपि च
शिवालयेषु चौदेशे पार्थिवार्चा विधीयते शुद्धप्रवेश सम्भूतां मृदमाहृत्य यत्तरः शिवलिङ्गं प्रकल्पेत सावधानतया द्विजाः विप्रे गौरा स्मृताशोना बाहुजे पीतवर्णका वैश्ये कृष्णापादजाते ह्यतवा यत्र वा भवेत् संगृह्य मृत्तिकां लिङ्गं निर्माणार्थं प्रयत्तरः अतीव शुभदेजे च स्थापयेत्तामृतं शुभां संशोभित जलेनापि पिण्डीकृत्य शनैः शनैः विधीयेत शुभं लिङ्गं पार्थिवं वेदमार्गदः ततः सम्पूजयेद्भक्त्या भक्तिमुक्ति फलाप्तये तत्प्रकारमहं वच्मि शृणुध्वं स विधानतः नमः शिवाय मन्त्रेण अर्चनद्रव्यं च प्रोक्षयेत् भूरसीदी च मन्त्रेण क्षेत्रसिद्धिं प्रकारयेत् आपोऽस्मान् इति मन्त्रेण जलसंस्कारमाचरेत् नमस्ते रुद्रमन्त्रेण फाटिकाबन्धमुच्यते शम्भवायेति मन्त्रेण क्षेत्रशुद्धिं प्रकारयेत् नमः पूर्वेण कुर्यात् पञ्चामृतस्यापि प्रोक्षणम् नीलग्रीवाय मन्त्रेण नमः पूर्वेण भक्तिमान् चरे शङ्करलिङ्गस्य प्रतिष्ठापनमुत्तमम् भक्तितस्तत एतत्ते रुद्रायेति च मन्त्रः आसनम् रमणीयम् वै दद्याद् वैदिकमार्गकृत् मानो महान्तमिति च मन्त्रेणावाहनम् चरेत् याते रुद्रेण मन्त्रेण सञ्चरेद् उपवेशनम् मन्त्रेण यामिषुमिति न्यासम् कुर्या शिवस्य च अभ्यवोचदिति प्रेर्णा प्रेम्णा अभिवासम् मनुनाचरेत् मनुनाजौ जीव इति देवतान्यासमाचरेत् असौ यो अवसर्पतीति चाचरेत् उपसर्पणम् नमोऽस्तु नीलग्रीवायेति पाद्यम् मनुनाहरेत् अर्घ्यम् च रुद्रगायत्र्या आचमनम् त्रयम्बकेन च पयः पृथिव्यामिति च पयसा स्नानमाचरेत् दधिक्रावण्येति मन्त्रेण धृति स्नानम् च कारयेत् घृते स्नानम् खलु घृतम् घृतायादेति मन्त्रतः मधुवादा मधुनक्तम् मधुमान्न इति त्रिचा मधुकण्ठस्नपनम् प्रोक्तम् इति पञ्चामृतम् स्मृतम् अथवा पाद्यमन्त्रेण स्नानपञ्चामृतेन च मानस्तोके इति प्रेम्णा मन्त्रेण कटिबन्धनम् नमो धृष्णवे इति वा उत्तरीयम् च धापयेत् यातेहेतिरिति प्रेम्णा ऋक्चतुष्केन वैदिकः शिवाय विधिना भक्तश्चरेत् वस्त्रसमर्पणम् नमश्वभ्य इति प्रेम्णा गन्धम् दद्यादृता सुधीः नमस्तक्षभ्य इति चाक्षतान् मन्त्रेण चार्पयेत् नमः पार्याय इति वा पुष्पम् मन्त्रेण चार्पयेत् नमः पर्ण्याय इति वा बिल्वपत्रसमर्पणम् नमः कपर्दिने चेति धूपम् दद्याद्यथाविधि दीपम् दद्याद्यथोक्तम् तु नम आशव इतृचा नमो ज्येष्ठाय मन्त्रेण दद्या नैवेद्यमुत्तमम् मनुनात्रेऽम्बकमिति पुनराचमनम् स्मृतम् इमा रुद्रायेति रुचा कुर्यात्फलसमर्पणम् नमो व्रज्यायेति रुचा सकलम् शम्भवे अर्पयेत् मानो महान्तमिति च मानस्तोके इति ततः मन्त्रद्वयेनैकादशाक्षतीर्रुद्रान् प्रपूजयेत् हिरण्यगर्भ इति वृता दक्षिणाम् हि समर्पयेत् देवस्यत्येति मन्त्रेण अभिषेकम् चरेद्भुतः दीपमन्त्रेण वाचम्भोर्नीराजनविधिश्चरेत् पुष्पाञ्जलिम् चरेद्भक्त्या इमा रुद्राय चतृचा मानो महान्तमिति च चरेत्प्राज्ञप्रदक्षिणाम् मानस्तोकेति मन्त्रेण साष्टाङ्गम् प्रणमे सुधीः एषते इति मन्त्रेण शिवमुद्राम् प्रदर्शयेत् यतो यत इत्यभयाम् ज्ञानाख्याम् त्र्यम्बकेन च नमः सेनेति मन्त्रेण महामुद्राम् प्रदर्शयेत् दर्शयेद्धेनुमुद्राम् च नमो गोभ्यरुचानयाम् पञ्चमुद्रा प्रदर्श्याथ शिवमन्त्रजपम् चरेत् शतरुद्रियमन्त्रेण जपेद्वेदविचक्षणः ततः पञ्चाङ्गपाठम् च कुर्याद्वेदविचक्षणः देवागासिति मन्त्रेण कुर्यात् शम्भोर्विसर्जनम् इत्युक्त शिवपूजाय व्यासतो वैदिको विधिः समासतश्च शृणुत वैदिकम् विधिमुत्तमम् रुचा सद्यो जातमिति मृदाहरणम् आचरेत् वामदेवाय इति च जलप्रक्षेपमाचरेत् अघोरेण च मन्त्रेण लिङ्गनिर्माणमाचरेत् तत्पुरुषाय मन्त्रेण आह्वानम् कुर्याद्यथाविधि संयोजयेत् वेदिकायाम् ईशानमनुनाहरम् अन्यत् सर्वं विधानं च कुर्यात् संक्षेपतः सुधीः पञ्चाक्षरेण मन्त्रेण गुरुदत्तेन वा तथा कुर्यात् पूजां षोडशोपचारेण विधिवत् सुधीः भवाय भवनाजाय महादेवाय धीमहि उग्राय उग्रनाजाय शर्वाय शशिमौलिने अनेन मनुना वापि पूजये शङ्करं सुधीः सुभक्त्या च भ्रमं त्यक्त्वा भक्तीव फलतः शिवः इत्यपि प्रोक्तमादृत्य वैदिकक्रमपूजनं प्रोचते अन्यविधिः सम्यक्
साधारणतया द्विजाः पूजा पार्थिवलिङ्गस्य सम्प्रोक्ता शिवनामभिः ता शृणुध्वं मुनिश्रेष्ठाः सर्वकामप्रदायिनीम् हरो महेश्वर शम्भुः शूलपाणिः पिनाकधृक् शिवः पशुपतिश्चैव महादेव इति क्रमाद् मृदाहरणसङ्घट्ट प्रतिष्ठाह्वानमेव च स्नपनं पूजनं चैव क्षमस्वेति विसर्जनम् ओङ्कारादिचतुर्थ्यन्तैर्नमोऽन्तैर्नामभिक्रमाद् कर्तव्या च क्रिया सर्वा भक्त्या परमया मुदा कृत्वान्यासविधिं सम्यक् षडङ्गं करयोस्तथा षडक्षरेण मन्त्रेण ततो ध्यानं समाचरेत् कैलासपीठासनमध्यसंस्थं भक्तः सनन्दादिभिरर्च्यमानं भक्तार्तिदावानरमप्रमेयं ध्यायेदुमालिङ्गित विश्वभूषणं ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् सुतम् अमरघनैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् इति ध्यात्वा च सम्पूज्य पार्थिवं लिङ्गमुत्तमं जपेत् पञ्चाक्षरं मन्त्रं गुरुदत्तं यथाविधि स्तुतिभिश्चैव देवेशं सुवीद प्रणमन् सुधीः नानाविधाभिर्विप्रेन्द्राः पठेद्वै शतरुद्रियं ततः साक्षत पुष्पाणि गृहीत्वाञ्जलिना मुदा प्रार्थये चङ्करं भक्त्या मन्त्रैरेभिः सुभक्तितः तावकस्त्वद्गुणप्राणस्त्वच्चित्तोऽहं सदा मृड कृपानिधे इति ज्ञात्वा भूतनाथ प्रसीद मे अज्ञानाद् यदि वा ज्ञानाजपं पूजादिकं मया कृतं तदस्तु सफलं कृपया तव शङ्कर अहं पापो महानद्य पावनश्च भवान् महान् इति विज्ञाय गौरीश यदिच्छसि तथा कुरु वेदैः पुराणैः सिद्धान्तैर्ऋषिभिर्विविधैरपि न ज्ञातोऽसि महादेव कुतोऽहं त्वां सदाशिव यथा तथा त्वदीयोऽस्मि सर्वभावैर्महेश्वर रक्षणीयस्त्वयाहं वै प्रसीद परमेश्वर इत्येवं चाक्षतान् पुष्पान्यारोप्य च शिवोपरि प्रणमेद्भक्तिदः शम्भुं साष्टाङ्गं विधिवन्मुने ततः प्रदक्षिणां कुर्यात् यथोक्तविधिना सुधीः पुनस्तुवीद देवेशं सुतिभिः श्रद्धयान्वितः ततो गलरवं कृत्वा प्रणमेत्सु विनम्रधीः कुर्याद्विज्ञप्तिमादृत्य विसर्जनमथाचरेत् इत्युक्ता मुनिशार्दूलाः पार्थिवार्चाविधानदः भुक्तिदा मुक्तिदा चैव शिवभक्तिविवर्धिनी इत्यध्यायं शुचिस्तेन यः पठे शृणुयादपि सर्वपापविशुद्धात्मा सर्वान् कामानवाप्नुयात् आयुरारोग्यदं चैव यशस्यं स्वर्ग्यमेव च पुत्रपौत्रादिसुखदम् आख्यानम् इदमुत्तमम् इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां साध्यसाधनखण्डे पार्थिवलिङ्गपूजा विधिवर्णनो नाम विंशोऽध्यायः ॐ ॐ अथ एकविंशोऽध्यायः कामना अनुरोधेन पूजने शिवलिङ्गसङ्ख्याभिधानम् ऋषयवूचुः सूतसूतमहाभागव्यासशिष्य नमोऽस्तु ते सम्यगुक्तं त्वया तात पार्थिवार्चाविधानकम् कामनाभेदमाश्रित्य सङ्ख्यां ब्रूहि विधानदः शिवपार्थिवलिङ्गानां कृपया दीनवत्सल सूत उवाच शृणुध्वं ऋढयः सर्वे पार्थिवार्चाविधानकम् यस्यानुष्ठानमात्रेण कृतकृत्यो भवेन्नरः अकृत्वा पार्थिवं लिङ्गं योऽन्यदेवं प्रपूजयेत् वृथा भवति सा पूजा दमदानादिकं वृथा सङ्ख्या पार्थिवलिङ्गानां यथा कामं निगद्यते सङ्ख्या सद्यो मुनिश्रेष्ठनिश्चयेन फलप्रदा प्रथमावाहनं तत्र प्रतिष्ठा पूजनं हृदक् लिङ्गाकारं समं तत्र सर्वं ज्ञेयं हृदक् हृदक् विद्यार्थीपुरुषः प्रीत्या सहस्रमितपार्थिवं पूजये शिवलिङ्गं तु निश्चयात्तत्फलप्रदं नरः पार्थिवलिङ्गानां धनार्थी च तदर्थकं पुत्रार्थी सार्धसाहस्रं वस्त्रार्थी शतपञ्चकं मोक्षार्थी कोटिगुणितं भूकामश्च सहस्रकं दयार्थी च त्रिसाहस्रं तीर्थार्थी द्विसहस्रकम् सुहृत्कामी त्रिसाहस्रं वश्यार्थी शतमष्टकं मारणार्थो शतशतं मोहनार्थी शताष्टकम् उच्चाटनपरश्चैव सहस्रं च यथोक्ततः स्तम्भनार्थी सहस्रं तु द्वेषनार्थी तदर्थकं निगडान्मुक्तिकामस्तु सहस्रं सार्धमुत्तमं महाराजभये पञ्चशतं ज्ञेयं विचक्षणैः चौरादिसङ्कटे ज्ञेयं पार्थिवानां शतद्वयं डाकिन्यादिभये पञ्चशतमुक्तं च पार्थिवम् दारिद्र्ये पञ्चसाहस्रमयुतं सर्वकामदम् अथ नित्यविधिं वक्ष्ये शृणुध्वं मुनिसत्तमाः
एकपापहरं प्रोक्तं द्विलिंगं एकं पापहरं प्रोक्तं द्विलिंगं चार्थसिद्धिदं त्रिलिंगं सर्वकामानां कारणं परमीरितं उत्तरोत्तरमेवं स्यात् पूर्वोक्त गणनावधि मतांतरमधो वक्ष्ये संख्यायां मुनिभेदतः लिंगानामयुतं कृत्वा पार्थिवानां सुबुद्धिमान् निर्भयो हि भवे नूनं महाराज भयं हरेद कारागृहादि मुक्त्यर्थं अयुतं कारयेद्बुधः डाकिन्यादिभये सप्तसहस्रं कारये तथा सहस्राणि पञ्चपञ्चाशद् अपुत्रस्तत्प्रकारयेत् लिङ्गानामयुतेनैव कन्यकासन्ततिं लभेत् लिङ्गानामयुतेनैव विश्वाद्यैश्वर्यमाप्नुयात् लिङ्गानां प्रयुतेनैव चतुलां श्रियमाप्नुयात् कोटिमेगां तु लिङ्गानां यः करोति नरो भवि शिव एव हि भवेत् सोऽपि नात्र कार्याविचारणा अर्चा पार्थिवलिङ्गानां कोटियज्ञफलप्रदा भुक्तिरा मुक्तिरा नित्यं दद कामार्थिनां नृणां विना लिङ्गाचनं यस्य कालो यच्छति नित्यजः महाहानिर्भवेत्तस्य दुर्वृत्तस्य दुरात्मनः एकतः सर्वदानानि व्रतानि विविधानि च तीर्थानि नियमा यज्ञा लिङ्गार्चा चैकतः स्मृता कलौ लिङ्गार्चनं श्रेष्ठं यथा लोके प्रदृश्यते तथान्यन्नास्ति शास्त्राणाम् एष सिद्धान्तनिश्चयः भुक्तिमुक्तिप्रदं लिङ्गं विधापन्निवारणं पूजयित्वा नरो नित्यं शिवसायुज्यमाप्नुयात् शिवनाममयं लिङ्गं नित्यं पूज्यं महर्षिभिः यतश्च सर्वालगे यतश्च सर्वलिङ्गेषु तस्मात् पूज्यं विधानतः उत्तमं मध्यमं नीचं त्रिविधं लिङ्गमीरितं मानतो मुनिशार्दूल तच्छृणुध्वं वदाम्यहं चतुरङ्गुलमुच्छ्रायं रम्यवेदिकयायुधम् उत्तमं लिङ्गमाख्यातं मुनिभिः शास्त्रकोविदैः तदर्थं मध्यमं प्रोक्तं तदर्थम् अधमं स्मृतम् इत्थं त्रिविधमाख्यातम् उत्तरोत्तरतः परम् अनेकलिङ्गं यो नित्यं भक्तिश्रद्धासमन्वितः पूजयेत् स लभेत् कामान् मनसा मानसेप्सितान् न लिङ्गाराधनात् अन्यत् पुण्यं वेदचतुष्टये विद्यते सर्वशास्त्राणाम् एष एव विनिश्चयः सर्वमेतत् परित्यज्य कर्मजालम् अधेषदः भक्त्या परमया विद्वान् लिङ्गमेकं प्रपूजयेत् लिङ्गेऽर्चितेऽर्चितं सर्वं जगत्स्थावरजङ्गमं संसाराम्भुरिमग्नानां नान्यत्तरणसाधनम् अज्ञानतिमिरान्धानां विषयासक्तचेतसां प्लवो नान्योऽसि जगति लिङ्गाराधनमन्तरा हरिब्रह्मादयो देवा मुनयो यक्षराक्षसाः गन्धर्वा चारणा सिद्धा दैतेया दानवा तथा नागासेज प्रभृतयो गरुडाद्याः खगा तथा सप्रजापतयश्चान्ये मनवः किन्नरा नराः पूजयित्वा महाभक्त्या लिङ्गं सर्वार्थसिद्धिदं प्राप्ता कामानभीष्टांश्च तांस्तान् सर्वान् हृदि स्थितान् ब्राह्मणक्षत्रियो वैश्यः शूद्रो वा प्रतिलोमदः पूजये सततं लिङ्गं तत्तन्मन्त्रेण सादरं किं बहूक्तेन मुनयः श्रीनामपि तथान्यदः अधिकारोऽसि सर्वेषां शिवलिङ्गार्चने द्विजाः द्विजानां वैदिकेनापि मार्गेणाराधनं वरम् अन्येषामपि जन्तूनां वैदिकेन न सम्मतं वैदिकानां द्विजानां च पूजा वैदिकमार्गदः कर्तव्या नान्यमार्गेण इत्याह भगवान् शिवः तथीची गौतमादीनां शापेनाधग्धचेतसां द्विजानां जायते श्रद्धा नैव वैदिककर्मणि यो वैदिकमनाधृत्य कर्मं स्मार्तमधापि वा अन्यत् समाचरेन्मर्त्यो सङ्कल्पफलं लभेत् इत्थं कृत्वार्चनं शम्भोर्नैवेद्यान्तं विधानत पूजयेत् अष्टमूर्तींश्च तत्रैव त्रिजगन्मयी स्थिरापो नलो वायुराकाशसूर्यसोमकौ यजमान इति त्वष्टौ मूर्तयः परिकीर्तिताः सर्वो भवश्च रुद्रश्च उग्रो भीम इतीश्वरः महादेवः पशुपतिरेतान्मूर्तिभिरर्चयेत् पूजयेत् परिवारं च ततः शम्भोः सुभक्तितः ईशानादिक्रमात्तत्र चन्दनाक्षत पत्रकैः ईशानं नन्दिनं चण्डं महाकालं च भृङ्गिनं वृषं स्कन्दं कपर्दीशं सोमं शुक्रं च तत्क्रमात् अग्रतो वीरभद्रं च पृष्ठे कीर्तिमुखं दधा तद एकादशान् रुद्रान् पूजयेद्विधिना ततः ततः पञ्चाक्षरं जप्त्वा शतरुद्रियमेव च सुतीर्णानाविधा कृत्वा पञ्चाङ्गपठनं तथा ततः प्रदक्षिणां कृत्वा नत्वा लिङ्गं विसर्जयेत् इति प्रोक्तमथेशं च शिवपूजनमादरात् रात्रावुदङ्मुखः कुर्यादेवकार्यं सदैव हि शिवार्चनं सदाप्येवं शुचिः कुर्यादुदङ्मुखः न प्राचीमघृतः शम्भोर्नोदीचीं चे शक्तिसंहितां न प्रतीचीं यतः पृष्टम् अतो ग्राह्यं समाश्रयेत्
विना भस्मत्रिपुण्ड्रेण विना रुद्राक्षमालया बिल्वपत्रं विना नैव पूजये शङ्करं बुधः भस्मा प्राप्तो मुनिश्रेष्ठः प्रवृत्ते शिवपूजने तस्मान् मृदापि कर्तव्यं ललाटे जत्रिपुण्ड्रकम् इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां साध्यसाधनखण्डे पार्थिवपूजनवर्णनं नाम एकविंशोऽध्यायः। ॐ ॐ अथ द्वाविंशोऽध्यायः शिवनैवेद्यभक्षणनिर्णयः बिल्वमाहात्म्यं च ऋषय ऊचुः अग्राह्यं शिवनैवेद्यम् इति पूर्वं श्रुतं वचः ब्रूही तन्निर्णयं बिल्वमाहात्म्यम् अपि सन्मुने सूत उवाच शृणुध्वं मुनयः सर्वे सावधानतयाधुना सर्वं वदामि सम्प्रीत्या धन्या योऽयं शिवव्रताः शिवभक्तशुचिः शुद्धः सद्व्रती दृढनिश्चयः भक्षे शिवनैवेद्यं त्यजेद् अग्राह्यभावनां दृष्ट्वापि शिवनैवेद्यं यान्ति पापानि दूरतः भुक्ते तु शिवनैवेद्ये पुण्यान्यायान्ति कोटिजः अलं यागसहस्रेणाप्यलं यागार्बुदैरपि भक्षिते शिवनैवेद्ये शिवसायुज्यमाप्नुयात् यद्गृहे शिवनैवेद्यप्रचारोऽपि प्रजायते तद्गृहं पावनं सर्वम् अन्यपावनकारणम् आगतं शिवनैवेद्यं गृहीत्वा शिरसा मुदा भक्षणीयं प्रयत्नेन शिवस्मरणपूर्वकम् आगतं शिवनैवेद्यम् अन्यदा ग्राह्यमित्यपि बिलवे पापसम्बन्धो भवत्येव हि मानवः न यस्य शिवनैवेद्यग्रहणेच्छा प्रजायते स पापिष्टगरिष्ठस्यान् नरकं यात्यपि ध्रुवं हृदये चन्द्रकान्ते च स्वर्णरूप्यादिनिर्मिते शिवदीक्षावता भक्तेनेदं भक्ष्यमिदीर्यते शिवदीक्षान्वितो भक्तो महाप्रसादसंज्ञकं सर्वेषामपि लिङ्गानां नैवेद्यं भक्षये शुभम् अन्यदीक्षायुतनृणां शिवभक्तिरदात्मनां शृणुध्वं निर्णयं प्रीत्या शिवनैवेद्यभक्षणे शालग्रामोद्भवे लिङ्गे रसलिङ्गे तथा द्विजाः पाषाणे राजते स्वर्णे सुरसिद्धप्रतिष्ठिते काश्मीरे स्फाटिके रत्ने ज्योतिर्लिङ्गेषु सर्वजः चान्द्रायण समं प्रोक्तं शम्भोर्नैवेद्यभक्षणं ब्रह्माऽपि शुचिर्भूत्वा निर्माल्यं यस्तु धारयेत् भक्षयित्वा धृतं तस्य सर्वपापं प्रणश्यति चण्डाधिकारो यत्रास्ति तद्भोक्तव्यं न मानवैः चण्डाधिकारो नो यत्र भोक्तव्यं तच्च भक्तितः बाणलिङ्गे च लोहे च सिद्धलिङ्गे स्वयंभुवि प्रतिमासु च सर्वासु न चण्डो अधिकृतो भवेत् स्नापयित्वा विधानेन यो लिङ्गस्नपनोदकं त्रिस्पिबेत् त्रिविधं पापं तस्येहाशु विनश्यति अग्राह्यं शिवनैवेद्यं पत्रं पुष्पं फलं जलं शालग्रामशिलासङ्गात् सर्वं याति पवित्रतां लिङ्गोपरिचयद्रव्यं तदग्राह्यं मुनीश्वरा सुपवित्रं च तज्ञेयं यल्लिङ्गस्पर्शभाषितः नैवेद्यनिर्णयः प्रोक्तम् इत्थं वो मुनिसत्तमाः शृणुध्वं बिल्वमाहात्म्यं सावधानतया दरात् महादेवस्वरूपोऽयं बिल्वो देवैरपि स्तुतः यथा कथञ्चिदेतस्य महिमा ज्ञायते कथं पुण्यतीर्थानि यावन्ति लोकेषु प्रतिदान्यपि तानि सर्वाणि तीर्थानि बिल्वमूले वसन्ति हि बिल्वमूले महादेवं लिङ्गरूपिणमव्ययम् यः पूजयति पुण्यात्मा स शिवं प्राप्नुयाध्रवं बिल्वमूले जलैर्यस्तु मूर्धानम् अभिचिञ्चति स सर्वतीर्थस्नातः स्यात् स एव भुवि पावनः एतस्य बिल्वमूलस्था मूलस्य अथालवालमनुत्तमं जलाकुलं महादेवो दृष्ट्वा तुष्टो भवत्यलं पूजयेद्बिल्वमूलं यो गन्धपुष्पादिभिर्नरः शिवलोकमवाप्नोति सन्ततिर्वर्धते सुखं बिल्वमूले दीपमालां यः कल्पयति सादरम् तत्त्वज्ञानसम्पन्नो महेशान्तर्गतो भवेद् बिल्वशाखां समादाय हस्तेन नवपल्लवं गृहीत्वा पूजयेद्बिल्वं स च पापैः प्रमुच्यते बिल्वमूले शिवरतं भोजयेद्यस्तु भक्तितः एकं वा कोटिगुणितं तस्य पुण्यं प्रजायते बिल्वमूले क्षीरयुक्तम् अन्नम् आज्येन संयुतं यो दद्या शिवभक्ताय स दरिद्रो न जायते साङ्गोपाङ्गमिति प्रोक्तं शिवलिङ्गप्रपूजनम् प्रवृत्तानां निवृत्तानां भेदतो द्विविधं द्विजाः प्रवृत्तानां पीठपूजा सर्वाभीष्टप्रदा भुवि पात्रेणैव प्रवृत्तस्तु सर्वपूजां समाचरेत् नैवेद्यमभिषेकान्ते शाल्यन्नेन समाचरेत् पूजान्ते स्थापये लिङ्गं पुटे शुद्धे पृथगृहे करपूजानिवृत्तानां स्वभोज्यं तु निवेदयेत् निवृत्तानां परं सूक्ष्मं लिङ्गमेव विशिष्यते विभूत्यभ्यर्चनं कुर्यात् विभूतिं च निवेदयेत् पूजां कृत्वा तथा लिङ्गं शिरसाधारयेत्सदा इति श्रीशिवमहापुराणे
प्रथमायां विद्येश्वर संहितायां साध्य साधन खंडे शिव नैवेद्य वर्णनो नाम द्वाविंशोऽध्यायः। ओम ओम अथ त्रयोविंशोऽध्यायः। रुद्राक्ष महात्म्यं शिव नाम महिमा च ऋषयवूजुः सूत सूत महाभाग व्यास शिष्य नमोस्तुते। तदेव व्यासतो ब्रूहि भस्ममाहात्म्यमुत्तमं तथा रुद्राक्षमाहात्म्यं नाम माहात्म्यमुत्तमं त्रितयं ब्रूहि सुप्रीत्या ममानन्दय मानसं। सूत उवाच साधु पृष्टं भवद्भिश्च लोकानां हितकारकं भवन्तो वै महाधन्याः पवित्राः कुलभूषणाः येषां चैव शिवः साक्षात् दैवतं परमं शुभं सदाशिवकथा लोके वल्लभा भवतां सदा। ते धन्या च कृतार्था च सफलं देहधारणम् उद्धृतं च कुलं तेषां ये शिवं समुपासते शिवनाम मुखे यस्य सदाशिव शिवेति च पापानि न स्पृशन्त्येव। खदिराङ्गारकं यथा श्रीशिवाय नमस्तुभ्यं मुखं व्याहरते यदा तन्मुखं पावनं तीर्थं सर्वपापविनाशनं तन्मुखं च ततः यो वै पश्यति प्रीतिमानरः तीर्थजन्यं फलं तस्य भवतीति सुनिश्चितम्। यत्र त्रयं सदा तिष्ठेत् एतच्छुभतरं द्विजाः तस्य स्पर्शनमात्रेण वेणी स्नानफलं लभेत् शिवनाम विभूतिश्च तथा रुद्राक्ष एव च। एतत्त्रयं महापुण्यं त्रिवेणी सदृशं स्मृतम् एतत्त्रयं शरीरे च यस्य तिष्ठति नित्यजः तस्यैव दर्शनं लोके दुर्लभं पापहारकं तद्दर्शनं यथा वेणी नोभयोरन्तरं मनाक् एवं यो न विजानाति न पापिष्ठो न संशयः विभूतिर्यस्य नोभाले नाङ्गे रुद्राक्षधारणं नास्यं शिवमयीवाणी सन्त्यजेद् अधमं यथा शैवं नाम यथा गङ्गा विभूतिर्यमुनामथा। रुद्राक्षं विधिना प्रोक्ता सर्वपापविनाशिनी शरीरे च त्रयं यस्य तत्फलं चैकतस्थितम् एकतो वेणिकायाश्च स्नानजं तु फलं बुधैः तदेव तुलितं पूर्वं ब्रह्मणा हिदकारिणा समानं चैव तज्जातं तस्माद्धार्यं सदा बुधैः तद्दिनं हि समारभ्य ब्रह्मविष्णादिभिः सुरैः धार्यते त्रितयं तच्च दर्शनात् पापहारकं ऋषयवूचुः। ईदृशं हि फलं प्रोक्तं नामादित्रितयोद्भवं तन्माहात्म्यं विशेषेण वक्तुम् अर्हति सुव्रत। सूत उवाच ऋषयो हि महाप्रज्ञः तच्छैवा ज्ञानिनां वराः तन्माहात्म्यं हि तद्भक्त्या श्रुणुतादरतो द्विजाः स गूढम् अपि शास्त्रेषु पुराणेषु सुविश्वपि भवत्स्नेहान्मया विप्राः प्रकाशः क्रियते अधुना कस्तत्त्रितयमाहात्म्यं सञ्जानाति द्विजोत्तमाः महेश्वरं विना सर्वं ब्रह्माण्डे सदसत्परं वच्म्यहं नाम माहात्म्यं यथा भक्तिसमासदः श्रुणुत प्रीतितो विप्राः सर्वपापहरं परं शिवेदि नाम दावाग्निर्महापातकपर्वताः भस्मीभवन्त्यनायासात् सत्यं सत्यं न संशयः। पापमूलानि दुःखानि विविधान्यपि शौनक शिवनामैकनश्यानि नान्पनश्यानि सर्वथा। पापमूलानि दुःखानि विविधान्यपि शौनक शिवनामैकनश्यानि नान्यनश्यानि सर्वथा। सवैदिकस्त पुण्यात्मा सधन्यस्त बुधो मदः शिवनाम जपासक्तो यो नित्यं भुवि मानवः। भवन्ति विविधा धर्मास्तेषां सद्यः फलोन्मुखाः येषां भवति विश्वादः शिवनाम जपे मुने पादकानि विनश्यन्ति यावन्ति शिवनामदः भुवि तावन्ति पापानि क्रियन्तेन नरैर्मुने ब्रह्महत्यादि पापानां राशीन प्रपितिमान्मुने शिवनाम धृतं प्रोक्तं नाशक्यखिलान्नरैः। शिवनामदरीं प्राप्य संसाराभिं दरन्ति ये संसारमूलपापानि तानि नश्यन्त्य संशयं संसारमूलभूतानां पादकानां महामुने शिवनामकुठारेण विनाशो जायते ध्रुवं शिवनामामृतं पेयं पापदावानलार्दितैः पापदावाग्नितप्तानां शान्तिस्तेन विना नहि। शिवेदि नाम पीयूष वर्षधारा परिप्लुताः संसार दव मध्येऽपि न शोचन्ति कदाचन शिवनाम्नि महद्भक्तिर्जाता येषां महात्मनां तद्विधानां तु सहसा मुक्तिर्भवति सर्वथा। अनेकजन्मभिर्येण तपस्तप्तं मुनीश्वर शिवनाम्नि भवेद्भक्तिः सर्वपापापहारिणी यस्यासाधारणी शम्भो नाम्नि भक्तिरखण्डितां तस्यैव मोक्षः सुलभो नान्यस्येति मतिर्मम कृत्वाप्यनेकपापानि शिवनामजपादरः।
सर्वपाप विनिर्मुक्तो भवत्येव न संशयः भवन्ति भस्मसाद् वृक्षा दवदग्धा यथा वने तथा धावन्ति दग्धानि पापानि शिवनामदः यो नित्यं भस्मपूतांगः शिवनाम जपादरः स तरत्येव संसारमघोरम् अभिशौनक ब्रह्मस्वहरणं कृत्वा हत्वापि ब्राह्मणान् बहून् न लिप्यते नरः पापैः शिवनाम जपादरः विलोक्य वेदानखिलान् शिवनाम जपः परः संसारतरणोपाय इति पूर्वैर्विनिश्चितम् किं बहुक्या मुनिश्रेष्ठाः श्लोकेनैकेन वच्म्यहम् शिवनाम्नो महिमानम् सर्वपापापहारणम् पापानां हरणं शम्भोर्नाम्नः शक्तिर्हि पावनीम् शक्नोति पादकम् तावत् कर्तुम् नापि नरः क्वचिद् शिवनाम प्रभावेन लेभे सद्गतिमुत्तमाम् इन्द्रद्युम्न नृपः पूर्वम् महापापयुतो मुने यथा काचिद्विजायोषा असौ मुने बहुपापिनि शिवनाम प्रभावेन लेभे सद्गतिमुत्तमाम् इत्युक्तम् नो इत्युक्तम् वो द्विजश्रेष्ठा नाम माहात्म्यमुत्तमम् शृणुध्वम् भस्ममाहात्म्यम् सर्वपावन पावनम् इति श्रीशिवमहापुराणे प्रथमायाम् विद्येश्वरसंहितायाम् साध्यसाधनखण्डे शिवनाम माहात्म्यवर्णनम् नाम त्रयोविंशोऽध्यायः। ओम् अथ चतुर्विंशोऽध्यायः भस्ममाहात्म्यम्। सूत उवाच विविधं भस्मसंप्रोक्तं सर्वमङ्गलदं परं तत्प्रकारमहं वक्ष्ये सावधानतया शृणु। एकं येयं महाभस्म द्वितीयं स्वल्पसंज्ञकं महाभस्म इति प्रोक्तं भस्मनानाविधं परं तद्भस्म त्रिविधं प्रोक्तं स्रौतं स्मार्तं च लौकिकं। भस्मैव स्वल्पसंज्ञं हि बहुधा परिकीर्तितं स्रौतं भस्म तथा स्मार्तं द्विजानामेव कीर्तितम्। अन्येषामपि सर्वेषाम् अपरं भस्मलौकिकम् धारणं मन्त्रतः प्रोक्तं द्विजानां मुनिपुङ्गवैः। केवलं धारणं ज्ञेयम् अन्येषां मन्त्रवर्जितम्। आग्नेयमुच्यते भस्म दग्धं गोमयसम्भवं तदपि द्रव्यमित्युक्तं त्रिपुण्ड्रस्य महामुने। अग्निहोत्रोदितं भस्म सङ्ग्राह्यं वा मनीषिभिः अन्ययज्ञोदितं वापि त्रिपुण्ड्रस्य च धारणे। अग्निरित्यादिभिर्मन्त्रीजाबालोपनिषद्गतैः सप्तभिर्धूलनं कार्यं भस्मना स जलेन च वर्णानामाश्रमानां च मन्त्रतो अमन्त्रतोऽपि च त्रिपुण्ड्रोद्धूलनं प्रोक्तं जाबालैरादरेण च भस्मनोद्धूलनं चैव यथा तिर्यक्त्रिपुण्ड्रकं प्रमादादपि मोक्षाति न त्यजेत् इति विश्रुतिः। शिवेन विष्णुना चैव यथा तिर्यक्त्रिपुण्ड्रकं उमादेवी च लक्ष्मीश्च वाचात्याभिश्च नित्यजः ब्राह्मणे क्षत्रियैर्वैश्यैः शूद्रैरपि च सङ्करैः अपभ्रंशैर्धृतं भस्म त्रिपुण्ड्रोद्धूलनात्मना। उद्धूलनं त्रिपुण्ड्रं च श्रद्धया नाचरन्ति ये तेषां नातिसमाचारो वर्णाश्रमसमन्वितः। उद्धूलनं त्रिपुण्ड्रं च श्रद्धया नाचरन्ति ये तेषां नातिविनिर्मुक्तिः संसारा जन्मकोटिभिः। उद्धूलनं त्रिपुण्ड्रं च श्रद्धया नाचरन्ति ये तेषां नातिशिवज्ञानं कल्पकोटिशतैरपि। उद्धूलनं त्रिपुण्ड्रं च श्रद्धया नाचरन्ति ये ते महापादकैर्युक्ता इति शास्त्रीयनिर्णयः। उद्धूलनं त्रिपुण्ड्रं च श्रद्धया नाचरन्ति ये तेषाम् आचरितं सर्वं विपरीतफलाय हि महापादकयुक्तानां जन्तूनां सर्वविद्विषां त्रिपुण्ड्रोद्धूलनद्वेषी जायते सुदृढं मुने। शिवाग्निकार्यं ह्यकृत्वा कुर्यात् त्रियायुषात्मवित् मुच्यते सर्वपापैस्तु स्पृष्टेन भस्मना नरः। सितेन भस्मना कुर्यात् त्रिसन्ध्यं यस्त्रिपुण्ड्रकं सर्वपापविनिर्मुक्तः शिवेन सह मोदते। सितेन भस्मना कुर्याल्ललाटे तु त्रिपुण्ड्रकं योऽसावनादिभूतानि लोकानाप्तो मृतो भवेत्। अकृत्वा भस्मना स्नानं न जपेद्वै षडक्षरं त्रिपुण्ड्रं च रचित्वा तु विधिना भस्मना जपेत्। अदयो वाधमो वापि सर्वपापान्वितोऽपि वा उषः पापान्वितो वापि मूर्खो वा पतितोऽपि वा यस्मिन् देशे वसेन्नित्यं भूतिशासनसंयुधः सर्वतीर्थैश्च कृतिभिः सान्निध्यं क्रियते सदा त्रिपुण्ड्रसहितो जीवः पूज्यः सर्वैः सुरासुरैः पापान्वितोऽपि शुद्धात्मा किं पुनः श्रद्धया युधः। यस्मिन् देशे शिवज्ञानी भूतिशासनसंयुधः गतो यदृच्छयाद्यापि तस्मिं स्तीर्थाः समागताः बहुनात्र किमुक्तेन धार्यं भस्मं सदा बुधैः लिङ्गार्चनं सदा कार्यं जप्यो मन्त्रश्च अक्षरः
ब्रह्मणा विष्णुना वापि रुद्रेण मुनिभिः सुरैः भस्मधारणमाहात्यं न शक्यं परिभाषितुम् इति वर्णाश्रमाचारो लुप्ता वर्णक्रियोऽपि च पापासकृत्त्रिपुण्ड्रस्य धारणात्स्वपि मुच्यते ये भस्मधारणं त्यक्त्वा कर्म कुर्वन्ति मानवाः तेषां नादिविनिर्मोक्षः संसाराज्जन्मकोटिभिः तेनाधीतं गुरोः सर्वं तेन सर्वमनुष्ठितं येन विप्रेण शिरसि त्रिपुण्ड्रं भस्मना कृतं ये भस्मधारिणं दृष्ट्वा तरा कुर्वन्ति ताडनं तेषां चण्डालतो जन्म ब्रह्मन्नूह्यं विपश्चिता मानस्तोकेन मन्त्रेण मन्त्रितं भस्मधारयेत् ब्राह्मणक्षत्रियश्चैव प्रोक्तेष्वङ्गेषु भक्तिमान् वैश्यत्र्यम्बकेनैव शूद्रः पञ्चाक्षरेण तु अन्यासां विधवा स्त्रीणां विधिः प्रोक्तश्च शूद्रवत् पञ्चब्रह्मादिमनुभिर्गृहस्थस्य विधीयते त्र्यम्बकेन मनुना विधिर्वै ब्रह्मचारिणः अघोरेनाथमनुना इति नस्थविधिस्पृदः यतिस्तु प्रणवेनैव त्रिपुण्ड्रादीनि कारयेत् अतिवर्णाश्रमी नित्यं शिवोऽहं भावनात् परात् शिवयोगी च नियतम् ईशानेनापि धारयेत् न त्याज्यं सर्ववर्णैश्च भस्मधारणमुत्तमम् अन्यैरपि यथा जीवैः तदेति शिवशासनम् भस्मस्नानेन यावन्तः कनास्वाङ्गे प्रतिष्ठिताः तावन्ति शिवलिङ्गानि ततौ धत्ते हि धारकः ब्राह्मणा क्षत्रिया वैश्याः शूद्राश्चापि च शङ्कराः त्रियोध विधवा बालाः प्राप्ताः पाखण्डिका तथा ब्रह्मचारी गृहीयवन्यः सन्न्यासीवाव्रती तथा नार्यो भस्मत्रिपुण्ड्राङ्का मुक्ता एव न संशयः ज्ञानाज्ञानधृतो वापि मन्निदः समो यथा ज्ञानाज्ञानधृतं भस्म पावये सकलं नरं नाश्नीया जलमन्नमल्पमिवि वा भस्माक्षधृत्या विना भुक्त्वा वादगृही विनी वनीपदीयतिर्वर्णी तथा शङ्करः नाश्नीया जलमन्नमल्पमपि वा भस्माक्षधृत्या विना भुक्त्वा वादगृही वनीपदीर्यतिर्वर्णी तथा शङ्करः येनोभं नरकं प्रयाति सतदा गायत्रिजापेन तत्वर्णानां दृयते स्तु मुख्यप्रणवा जापेन मुक्तिर्भवेद् त्रिपुण्ड्रं ये विनिन्दन्ति निन्दन्ति शिवमेव ते धारयन्ति च ये भक्त्या धारयन्ति तमेव ते धिग्भस्मरहितं भालं धिग्भ्रामम् अशिवालयं धिग् अनीशार्चनं भन्म जन्म धिग्विद्याम् अशिवाश्रयां धिग्भस्मरहितं भालं धिग्भ्रामम् अशिवालयं धिगनीशार्चनं जन्म धिग्विद्याम् अशिवाश्रयां ये निन्दन्ति महेश्वरं त्रिजगताम् आधारभूतं हरं ये निन्दन्ति त्रिपुण्ड्रधारणकरं दोषस्तु तद्दर्शने ते वै शङ्करसूकरा सुरखर श्वक्रोष्टुकीटोपमा जाता एव भवन्ति पापपरमास्ते नारकाः केवलं ते दृष्ट्वा शशिभास्करौ निशिदिने स्वप्नेऽपि नो केवलं पश्यन्तु श्रीरुद्रसूक्तजपतो मुच्येत तेनाधृताः तत्सम्भाषणतो भवेद्भिनरकं निस्तारवानाचितम् ये भस्मादिविधारणं हि पुरुषं निन्दन्ति मन्दाहिते न तान्त्रिकस्त्वधिकृतो नोढ्वपुण्ड्रधरो मुने सन्तप्तचक्रचिह्नोऽत्र शिवयज्ञे बहिष्कृतः तत्रैते बहवो लोका बृहज्जा बालचोदिताः ते विचार्याः प्रयत्नेन ततो भस्मरतो भवेत् यच्चन्दनैश्चन्दनपिमिश्रं धार्यं हि भस्मैव त्रिपुण्ड्रभस्मना विभूतिभालोपदि किञ्चनापि धार्यं सदा नो यदि सन्ति बुद्धयः त्रिभित्रिपुण्ड्रमलकावधिधारणीयं भस्मद्विजाधिविरतो विधवाभिरेवं तद्वत्सदाश्रमभदां विशदा विभूतिर्धार्यापवर्गफलदां सकलाघहन्त्रीं त्रिपुण्ड्रं गुरुदेयस्तु भस्मना विधिपूर्वकं महापादकसङ्घातैर्मुच्यते च उपपादकैः ब्रह्मचारी गृहस्थो वा वानप्रस्थोऽथवा यतिः ब्रह्मक्षत्रा च विच्छूद्रा तथान्ये पतिताधमाः उद्धूलनं त्रिपुण्ड्रं च धृत्वा शुद्धा भवन्ति च भस्मनो विधिना सम्यक् पापराशिं विहाय च भस्मधारी विशेषेण श्रीगोहत्यादिपादकैः विरहत्याश्वहत्याभ्यां मुच्यते नात्र संशयः परद्रव्यापहरणं परदाराभिमर्शनं परनिन्दा परक्षेत्रहरणं परपीडनं सस्यारामादिहरणं गृहदावाहि कर्म च गोहिरण्य महिष्यादि तिलकम्बलवाससाम् अन्नधान्यजलादीनां नीचेभ्यश्च परिग्रह दाशवेश्यामतङ्गीषु वृषलीषु नटीषु च रजस्वलासुकन्यासु विधवासु च मैथुनं मांसचर्मरसादीनां लवणस्य च विक्रयः पैशून्यं कूटवादश्च साक्षिमित्याभिलाषिणाम् एवमादीन्यसङ्ख्यानि
पापानि विविधानि च सद्य एव विनश्यन्ति त्रिपुण्ड्रस्य च धारणात् शिवद्रव्यापहरणं शिवनिन्दां च कुत्रचित् निन्दा च विभक्तानां प्रायश्चित्तेन शुध्यति रुद्राक्षं यस्य गात्रेषु ललाटे तु त्रिपुण्ड्रकं चाण्डालोऽपि सम्पूज्यो वर्णवर्णोत्तमोत्तमः यानि तीर्थानि लोकेऽस्मिन् गङ्गाद्याः सरितश्च याः स्नातो भवति सर्वत्र ललाटे तु त्रिपुण्ड्रकं सप्तकोटिमहामन्त्राः पञ्चाक्षरपुरःसराः तथान्ये कोटिशो मन्त्राः शैव कैवल्यहेतवः अन्ये मन्त्रा च देवानां सर्वसौख्यकरा मुने ते सर्वे तस्य वश्या स्युर्यो बिभर्ति त्रिपुण्ड्रकं सहस्रं पूर्वजातानां सहस्रं जनयिष्यतां वंशजानां जातीनाम् उद्धरेत् यस्त्रिपुण्ड्रकृत् यः भुक्त्वा किलान् भोगान् दीर्घायुर्व्याधिवर्जितः जीवितान्ते च मरणं सुखेनैव प्रपद्यते अष्टैश्वर्यगुणोपेतं प्राप्य दिव्यवपुः शिवं दिव्यं विमानमारुह्य दिव्य त्रिदश सेवितं विद्याधराणां सर्वेषां गन्धर्वाणामहौजताम् इन्द्रादिलोकपालानां लोकेषु च यथाक्रमं भुक्त्वा भोगान् च विपुलान् प्रदेशानां पदेषु च ब्रह्मणः पदमासाद्य तत्र कन्या शतं रमेत् तत्र ब्रह्मायुषोमानं भुक्त्वा भोगाननेकजः विष्णुर्लोके लभेद्भोगं यावद्ब्रह्मशतान्यतः यावद्ब्रह्म शतात्ययः शिवलोकं ततः प्राप्य लब्ध्वेष्टं काममक्षयं शिवसायुज्यमाप्नोति संशयो नात्र जायतां सर्वोपनिषदां सारं समालोक्य मुहुर्मुहुः इदमेव हि निर्णीतं परं श्रेयस्त्रिपुण्ड्रकं विभूतिं निन्दते यो वै ब्राह्मणः सोऽन्यजातकः प्रयाति नरके घोरे यावद्ब्रह्मा च धर्मुखः श्राद्धे यज्ञे जपे होमे वैश्वदेवे सुरार्चने धृतत्रिपुण्ड्रः पूतात्मा मृत्युं जयति मानवः जलस्नानं मलत्यागे भस्मस्नानं सदा शुचि मन्त्रस्नानं हरेत् पापं ज्ञानस्नाने परं पदं सर्वतीर्थेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति भस्मस्नानकरो नरः भस्मस्नानं परं तीर्थं गङ्गास्नानं दिने दिने भस्मरूपी शिवः साक्षात् भस्मत्रैलोक्यपावनं न तदूनं न तद्ध्यानं न तद्दानं जपो न स त्रिपुण्ड्रेण विनायेन विप्रेण यदनुष्ठितम् वानप्रस्थस्य कन्यानां दीक्षादीननृणां तथा मध्याह्नः प्राग्जलैर्युक्तं परतो जलवर्जितम् एवं त्रिपुण्ड्रं यः कुर्यान् नित्यं नियतमानदः शिवभक्तस्य विज्ञेयो भुक्तिं मुक्तिं च विन्दति यत्यागेनैव रुद्राक्षम् एकोऽपि बहुपुण्यदः तस्य जन्म निरर्थं स्यात् त्रिपुण्ड्ररहितो यदि यस्याङ्गेनैव रुद्राक्षम् एकोऽपि बहुपुण्यदः तस्य जन्म निरर्थं स्यात् त्रिपुण्ड्ररहितो यदि एवं त्रिपुण्ड्रमाहात्यं समाधाकथितं मया रहस्यं सर्वजन्तूनां गोपनीयमिदं त्वया तिस्रो रेखा भवन्त्येव स्थानेषु मुनिपुङ्गवाः ललाटादिषु सर्वेषु यथोक्तेषु पुधैर्मुने भ्रुवोर्मध्यं समारभ्य यावदन्तो भवेद्भ्रुवोः तावत्प्रमाणं सन्धार्यं ललाटे च त्रिपुण्ड्रकम् मध्यमानामिकाङ्गुल्या मध्ये तु प्रतिलोमतः अङ्गुष्ठेन कृता रेखा त्रिपुण्ड्राख्याभिधीयते मध्येऽङ्गुलिभिरादाय तितिर्भिर्भस्मयत्तदः त्रिपुण्ड्रं धारयेद्भक्त्या भुक्तिमुक्तिप्रदं परं तिसॄणाम् अपि रेखानां प्रत्येकं नवदेवताः सर्वगात्रेषु सर्वत्राङ्गेषु तावक्ष्ये सावधानतया शृणु अकारो गार्हपत्याभिर्भूर्धर्मश्च रजो गुणः ऋग्वेदश्च क्रियाशक्तिः प्रातःसवनमेव च महादेवश्च रेखायाः प्रथमायाश्च देवता विज्ञेया मुनिशार्दूलः शिवदीक्षापरायणैः उकारो दक्षिणाग्निश्च नभस्तत्त्वं यजुस्तथा मध्यन्धिनं च सवनम् इच्छाशक्त्यन्तरात्मको महेश्वरश्च रेखाया द्वितीयायाश्च देवता विज्ञेया मुनिशार्दूलशिवदीक्षापरायणैः नकारा आह्वनीयौ च परमात्मा तमो दिवौ ज्ञानशक्तिस्सामवेदस्तृतीयं सवनं तथा शिवश्चैव स रेखाया तृतीयायाश्च देवता विज्ञेया मुनिशार्दूल शिवदीक्षापरायणैः एवं नित्यं नमस्कृत्य सद्भक्त्या स्थानदेवताः त्रिपुण्ड्रं धारये शुद्धौ भुक्तिमुक्तिं च विन्दति इत्युक्ता स्थानदेवाश्च सर्वाङ्गेषु मुनीश्वरः तेषां सम्बन्धिनो भक्त्या स्थानानि शृणु साम्प्रतं द्वात्रिंशत्स्थानके वार्धषोडशस्थानकेऽपि च अष्टस्थाने तथा चैव पञ्चस्थानेऽपि तान्यसेत्
उत्तमांगे ललाटे च कर्णयोर्नेत्रयोस्तथा नासावक्त्रगलेष्वेकम् हस्तयोरुभयोस्ततः कूर्परे मणिबन्धे च हृदये पार्श्वयोर्द्वयोः नाभौ मुष्कद्वये चैव मूर्वोर्गुल्फे च जानुनी जङ्घाद्वये पदद्वन्द्वे द्वात्रिंशत्स्थानमुत्तमम् अग्न्यभूवायुदिग्धे च दिक्पालान्वसुभिः सह धरा ध्रुवश्च सोमश्च आपश्चैवानिलोनलः प्रत्यूषश्च प्रभासश्च वसवोऽष्टौ प्रकीर्तिताः एतेषां नाम मात्रेण त्रिपुण्ड्रं धारयेद्भुतः कुर्याद्वा षोडशस्थाने त्रिपुण्ड्रं तु समाहितः शीर्षके च ललाटे च कण्ठे चांसद्वये भुजे कूर्परे मणिबन्धे च हृदये नाभिकर्षके पृष्ठे चैव प्रतिष्ठाय यजेत् तत्राश्विदैवते शिवं शक्तिं तथा रुद्रम् ईशं नारदमेव च वामादिरवशक्तिश्च एता षोडश देवताः नासत्यो दशरकश्चैव अश्विनौ द्वौ प्रकीर्तितौ अथवा मूर्ध्नीकेचे च कर्णयोर्वदने तथा बाहुद्वये च हृदये नाभ्याम् ऊर्युगे तथा जानुद्वये च पदयोः पृष्ठभागे च षोडश शिवश्चन्द्रश्च रुद्रः को विघ्नेशो विष्णुरेव वा श्रीश्चैव हृदये शम्भुस्तथा नाभौ प्रजापतिः नागश्च नागकन्याश्च उभयोर्ऋषिकन्यकाः पादयोश्च समुद्राश्च तीर्थाः पृष्ठे विशारदः इत्येवं षोडशस्थानम् अष्टस्थानमथोच्यते गुह्यस्थानं ललाटश्च कर्णद्वयमनुत्तमम् अंसयुग्मं च हृदयं नाभिरित्येवमष्टकम् ब्रह्मा च ऋषयः सप्त देवता च प्रकीर्तिताः इत्येवं तु समुद्दिष्टं भस्मविद्भिर्मुनीश्वराः अथवा मस्तकं बाहु हृदयं नाभिरेव च पञ्चस्थानान्यसु अमून्याहुर्धारणे भस्मवद्विज्जनाः यथासम्भवनं कुर्यात् देशकालाद्यपेक्षया उद्धुरणेऽपि शक्तश्चेत् त्रिपुण्ड्रादीनि कारयेत् त्रिनेत्रं त्रिगुणाधारं त्रिदेवजनकं शिवं स्मरन्नमः शिवायेति ललाटे तु त्रिपुण्ड्रकम् ईशाभ्यां नमेत्युक्त्वा पार्श्वयोश्च त्रिपुण्ड्रकम् बीजाभ्यां नमेत्युक्त्वा धारयेतु प्रकोष्ठयोः कुर्याद् अधः पितृभ्यां च उमेशाभ्यां तथोपरि भीमायेति ततः पृष्ठे शिरसः पश्चिमे तथा इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां भस्मधारणवर्णनो नाम चतुर्विंशोऽध्यायः ॐ ॐ अथ पञ्चविंशोऽध्यायः रुद्राक्षमाहात्म्यं सूत उवाच शौनकर्षे महाप्राज्ञ शिवरूपमहामते ऋणुरुद्राक्षमाहात्म्यं समासात् कथयाम्यहं शिवप्रियतमो ज्ञेयो रुद्राक्षः परपावनः दर्शनात् स्पर्शनाज्जाप्यात् सर्वपापहरस्मृदः पुरा रुद्राक्षमहिमा देव्यग्रे खदितो मुने लोकोपकरणार्थाय शिवेन परमात्मना शिव उवाच श्रूयतां तु महेशानि रुद्राक्षमहिमा शिवे कथयामि तव प्रीत्या भक्तानां हितकाम्यया दिव्यवर्षसहस्राणि महेशानि पुनः पुरा तपः प्रकुर्वतस्त्रस्तं मनः संयम्य वै मम स्वतन्त्रेण परेशेन लोकोपकृतिकारिणा लीलया परमेशानि चक्षुरुन्मीलितं मया पुटाभ्यां चारुचक्षुर्भ्यो पतिता जलबिन्दवः तत्राश्रुबिन्दुतो जाता वृक्षा रुद्राक्षसंज्ञकाः स्थावरत्वम् अनुप्राप्य भक्तानुग्रहकारणात् ते दत्ता विष्णुभक्तेभ्यश्चतुर्वर्णेभ्य एव च भूमौ गौडाद्भवांश्चक्रे रुद्राक्षा शिववल्लभान् मथुरायाम् अयोध्यायां लङ्कायामलये तथा सख्यादौ च तथा काश्यां देशेष्वन्येषु वा तथा परारसख्यपापौघ भेदनाच्युद्धिनोदनान् ब्राह्मणा क्षत्रिया वैश्याः शूद्रा जाता ममाज्ञयां रुद्राक्षास्ते पृथिव्यां तु तज्जातीयाः शुभाक्षकाः श्वेतरक्ताः पीतकृष्णा वर्णाज्ञेयाक्रमाद्बुधैः त्वजातीयं निर्धिर्धार्यं रुद्राक्षं वर्णदक्रमात् वर्णैः तत्फलं धार्यं भुक्तिमुक्तिफलेप्सुभिः शिवभक्तैर्विशेषेण शिवयोः प्रीतये सदा धात्रीफलप्रमाणं यत् श्रेष्ठमेतमुदाहृतं बदरीफलमात्रं तु मध्यमं सम्प्रकीर्तितम् अधमं च न मात्रं स्यात् प्रक्रियैषा परोच्यते शृणु पार्वति सुप्रीत्या भक्तानां हितकाम्यया बदरीफलमात्रं च यत् स्यात् किल महेश्वरी तथापि फलदं लोके सुखसौभाग्यवर्धनं धात्रीफलसमं यत् स्यात् सर्वादिष्टविनाशनं गुञ्जया सदृशं यत् स्यात् सर्वार्थफलसाधनं यथा यथा लघु स्यादि तथाधिकफलप्रदः एकैकतः फलं प्रोक्तं दशांशैरधिकं बुधैः
रुद्राक्षधारणं प्रोक्तं पापनाशन हेतवे तस्मा च धारणीयो वै सर्वार्थ साधनो ध्रुवं यथा च दृश्यते लोके रुद्राक्षः फलदः शुभः तथा दृश्यते न्या च मालिका परमेश्वरी समास्निग्धा दृढा स्थूला कंटकैः संयुता शुभाः रुद्राक्षाः कामदा देवी भुक्ति मुक्ति प्रदा सदा कृमिदुष्टं छिन्न भिन्नं कंटकैर्हीनमेव च प्रणयुक्तमवृत्तं च रुद्राक्षान् षड्विवर्जयेद् स्वयमेव कृतद्वारं रुद्राक्षं स्यादिहोत्तमं यत्तु पौरुषयत्नेन कृतं तन्मध्यमं भवेद् रुद्राक्षधारणं प्रोक्तं महापादकनाशनं रुद्र संख्याशतं धृत्वा रुद्ररूपो भवेन्नरः एकादश तपानीह धृत्वा यत्फलमाप्यते तत्फलं शक्यते नैव वक्तुं वर्षशतैरपि शतार्धेन युधैः पञ्चशतैर्वै मुकुटं मदं रुद्राक्षैर्विरचेत् सम्यक् भक्तिमान् पुरुषो नरः त्रिभिश्च तैः षष्टियुक्तैः स्त्रिरावृत्या तथा पुनः रुद्राक्षैरुपवीतं च निर्मीयाद् भक्तितत्परः शिखायां च त्रयं प्रोक्तं रुद्राक्षानामहेश्वरी कर्णयो षट् षट्चैव वामदक्षिणयो तथा शतमेकोत्तरं कण्ठे बाहो वै रुद्रसंख्ययां कूर्परद्वारयोस्तत्र मणिबन्धे तथा पुनः उपवीते त्रयं धार्यं शिवभक्तिरतैर्नरैः तेषानुवरितान् पञ्च संहितान् धारयेत् कटौ एतत्सङ्ख्याधृता येन रुद्राक्षाः परमेश्वरी तद्रूपं तु प्रणम्यति स्तुत्यं सर्वैर्महेश्वरम् एवं भोदं स्थितं ध्याने यदा कृत्वा तने जनं शिवेति व्याहरं चैव दृष्ट्वा पापैः प्रमुच्यते शताधिकसहस्रस्य विधिरेष प्रकीर्तितः तदभावे प्रकारोऽन्यः शुभः सम्प्रोच्यते मया शिखायाम् एकरुद्राक्षं शिरसा त्रिशतं वहेद् पञ्चाशच्च गले दध्यात् बाहोः षोडश षोडश मणिबन्धे द्वादश द्विस्कन्धे पञ्चशतं वहेत् अष्टोदशतैर्माल्यम् उपवीतं प्रकल्पयेत् एवं सहस्ररुद्राक्षं धारयेत् यो दृढव्रतः तं नमन्ति सुरा सर्वे यथा रुद्रस्तथैव सः एकं शिखायां रुद्राक्षं चत्वारिंशन् तु भस्तके द्वात्रिंशत्कण्ठदेशे तु वक्षस्यष्टोत्तरं शतम् एकैकं कर्णयो षट्षड् बाहो षोडश षोडश करयोर्विमानेन द्विगुणेन मुनीश्वर सङ्ख्या प्रीतिभृता येन सोऽपि शैव जनः परः शिववत्पूजनीयो हि वन्द्यः सर्वैरभीक्षशः शिरमीशानमन्त्रेण कर्णे तत्पुरुषेण च अघोरेण गले धार्यं तेनैव हृदयेऽपि च अघोरबीजमन्त्रेण करयो धारये सुधीः पञ्चदशाक्षघृतितां वामदेवेन चोदरे पञ्चब्रह्मविरङ्गैश्च त्रिमालां पञ्चसप्त च अथवा मूलमन्त्रेण सर्वानक्षांसु धारयेत् मद्यं मांसं तु लशुनं पलाण्डुं शीघ्रमेव च श्लेष्मान्तकं विद्वराहं भक्षणे वर्जये ततः वलक्षं रुद्राक्षं द्विजतनुभिरेवेह विहितं सुरक्तं क्षत्राणां प्रमुदितमुमे पीतमसकृत् ततो वैश्यैर्धार्यं प्रतिदिवसमावश्यकमहो तथा कृष्णं शूद्रैः हृदिगदितमार्गोऽयमगजे वर्णीवनि गृहपतिर्नियमेन दध्यात् एतद्रहस्यं परमो न हि जात तिष्ठेत् रुद्राक्षधारणमिदं सुकृतैश्च लभ्यं त्यक्वेदमेतत् अखिलान्नरकान् प्रयाति आदावामलकास्ततो लघुतरा रुग्णाददक्कण्टकैः सन्दष्टाः कृभिस्तनूपकरणत् छिद्रेण हीना तथा धार्यानैव शुभेप्सुभिश्चनकवद् रुद्राक्षमप्यं ततो रुद्राक्षमलिङ्गमङ्गलमुमे सूक्ष्मं प्रशस्तं सदा सर्वाश्रमानां वर्णानां स्त्रीशूद्राणां शिवाज्ञया धार्या सदैव रुद्राक्ष यतीनां प्रणवेन हि दिवा बिभ्रद्रात्रिकृतैः रात्रौ बिभ्रद्दिवा कृतैः प्रातर्मध्याह्नसायाह्ने मुच्यते सर्वपादकैः ये त्रिपुण्ड्रधरा लोके जटाधारिण एव ये रुद्राक्षधरास्ते वै यमलोकं प्रयान्ति न रुद्राक्षमेकं शिरसा बिभर्ति तथा त्रिपुण्ड्रं च ललाटमध्ये पञ्चाक्षरं ये हि जपन्ति मन्त्रं पूज्या भवद्भिः खलु देहि साधवः यस्याङ्गे नाति रुद्राक्षस्त्रिपुण्ड्रं भालपट्टके मुखे पञ्चाक्षरं नास्ति तमानयजमालयं ज्ञात्वा ज्ञात्वा तत्प्रभावं भस्म रुद्राक्षधारिणः ते पूज्या सर्वदास्माकं नोनेतव्या कदाचन एवम् आज्ञापयामास कालोऽपि निजकिङ्करान् तथेति मत्वा ते सर्वे तूष्णीमासन् सुविस्मिताः अत एव महादेवी रुद्राक्षोऽप्यघनाशनः तद्धरो मत्प्रियः शुद्धो यघवानपि पार्वती हस्ते बाहौ तथा मूर्ध्नि
रुद्राक्षं धारयेत्तु यः अवध्यः सर्वभूतानां रुद्ररूपी च रेद्भुवि सुरासुरानां सर्वेषां वन्दनीय सदा स वै पूजनीयो हि दृष्टस्य पापः च यथा शिवः ध्यानज्ञानावमुक्तोऽपि रुद्राक्षं धारयेत्तु यः सर्वपापविनिर्मुक्तः स याति परमां गतिं रुद्राक्षेण जपन् मन्त्रं पुण्यं कोटिगुणं भवेद् दशकोटिगुणं पुण्यं धारणाल्लभते नरः यावत्कालं हि जीवस्य शरीरस्तु भवेत् स वै तावत्कालं स्वल्पमूर्त्युर्न तं देवी विबाधते त्रिपुण्ड्रेण च संयुक्तं रुद्राक्षाविलसाङ्गकं मृत्युञ्जयं जपन्तं च दृष्ट्वा रुद्रफलं लभेत् पञ्चदेवप्रियश्चैव सर्वदेवप्रियस्तथा सर्वमन्त्राञ्जपेन्भक्तो रुद्राक्षमालया प्रिये विष्णादिदेवभक्ताश्च धारयेयुर्न संशयः रुद्रभक्तो विशेषेण रुद्राक्षान् धारये सदा रुद्राक्षविविधा प्रोक्तास्तेषान् भेदान् वदाम्यहम् शृणु पार्वती सद्भक्त्या भुक्तिमुक्तिफलप्रदान् एकवक्त्रशिवः साक्षाद् भुक्तिमुक्तिफलप्रदः तस्य दर्शनमात्रेण ब्रह्महत्याम्यपोहति यत्र सम्पूजितस्तत्र लक्ष्मीर्दूरतरा नहि नश्यन्त्युपद्रवाः सर्वे सर्वकामा भवन्ति हि विवक्त्रो देवदेवेशः सर्वकामफलप्रदः विशेषतः स रुद्राक्षो गोवधं नाशयेद्भुतं धृतं त्रिवक्त्रो यो हि रुद्राक्षः साक्षासाधनतः सदा तत्प्रभावाद् भवेयुर्वै विद्याः सर्वाः प्रतिष्ठिताः चतुर्वक्त्र स्वयं ब्रह्म नरहत्याम्यबोहति दर्शनास्पर्शनात् सद्यश्चतुर्वर्गफलप्रदः पञ्चवक्त्र स्वयं रुद्रः कालाद्निर्नामतः प्रभुः सर्वभुक्ति सर्वमुक्तिप्रदश्चैव सर्वकामफलप्रदः अगम्यागमनं पापम् अभक्ष्यसि च भक्षणम् इत्यादि सर्वपापानि पञ्चवक्त्रो व्यपोहति षड्वक्त्रः कार्तिकेयस्तु धारणा दक्षिणे भुजे ब्रह्महत्यादिकैः पापैर्मुच्यते नात्र संशयः सप्तवक्त्रो महेशानि ह्यनङ्गो नाम नामदः धारणा तस्य देवेशी दरिद्रो अपीश्वरो भवेत् रुद्राक्षश्चाष्टवक्त्रश्च वसुमूर्तिश्च भैरवः धारणा तस्य पूर्णायुर्मृतो भवति शूलभृत् भैरवो नववक्त्रश्च कपिलश्च मुनिस्मृतः दुर्गा वा अभीष्टात्री नवरूपा महेश्वरी तं धारयेद्वामहस्ते रुद्राक्षं भक्तिमत्परः सर्वेश्वरो भवेन्नूनं अमतुल्यो न संशयः दशवक्त्रो महेशानि स्वयं देवो जनार्दनः धारणा तस्य देवेशी सर्वान् कामानवाप्नुयात् एकादशमुखो यस्तु रुद्राक्षः परमेश्वरी सरुद्रो धारणा तस्य सर्वत्र विजयी भवेत् द्वादशास्यं तु रुद्राक्षं धारयेत् केशदेशके आदित्याश्चैव ते सर्वे द्वादशैव स्थिताश्चथा त्रयोदशमुखो विश्वे देवस्तद्धारणानरः सर्वान् कामानवाप्नोति सौभाग्यमङ्गलं लभेत् चतुर्दशमुखो यो हि रुद्राक्षः परमशिवः धारयेन्मूर्धितं भक्त्या सर्वपापं प्रणश्यति इति रुद्राक्षभेदा हि प्रोक्ता वै सुखभेदतः तत्तन् इति रुद्राक्षभेदा हि प्रोक्ता वै मुखभेदतः तत्तन्मन्त्रान् शृणु प्रीत्या क्रमाचैलेश्वरात्मजे ॐ ह्रीं नमः ॐ नमः क्लीं नमः ॐ ह्रीं नमः ॐ ह्रीं नमः ॐ ह्रीं हूं नमः ॐ हूं नमः ॐ हूं नमः ॐ ह्रीं हूं नमः ॐ ह्रीं नमः ॐ ह्रीं हूं नमः ॐ क्रौं क्षौं रौं नमः ॐ ह्रीं नमः ॐ नमः भक्तिश्रद्धायुधश्चैव सर्वकामार्थसिद्धये रुद्राक्षान् धारयेन्मन्त्रैर्देवानालस्य वर्जितः विना मन्त्रेण यो धत्ते रुद्राक्षं भुवि मानवः सयाति नरकं घोरं यावदिन्द्रा च दुर्दशं रुद्राक्षमालिनं दृष्ट्वा भूतप्रेतपिशाचकाः डाकिनी शाकिनी चैव ये चान्ये द्रोहकारकाः कृत्रिमं चैव यत्किञ्चित् अभिचारादिकं च यत् तत्सर्वं दूरतो याति दृष्ट्वा शङ्कितविग्रहं रुद्राक्षमालिनं दृष्ट्वा शिवो विष्णुः प्रसीदति देवी गणपतिः सूर्यः सुराश्चान्येऽपि पार्वती एवं ज्ञात्वा तु माहात्म्यं रुद्राक्षस्य महेश्वरी सम्यग्धार्या समन्त्राश्च भक्त्या धर्मविवृद्धये इत्युक्तं गिरिजाग्रेहि शिवेन परमात्मना भस्मरुद्राक्षमाहात्म्यं भुक्तिमुक्तिफलप्रदं शिवस्यादिप्रियो ज्ञेयौ भस्मरुद्राक्षधारिणौ तद्धारणप्रभावाभि भुक्तिर्मुक्तिर्न संशयः भस्मरुद्राक्षधारीयः शिवभक्तः स उच्यते पञ्चाक्षरजपासक्तः परिपूर्णश्च सन्मुखे विना भस्मत्रिपुण्ड्रेण विना रुद्राक्षमालया
पूजितोपि महादेवो नाभीष्टफलदायकः तत्सर्वं च समाख्यातं यत्पृष्टं हि मुनीश्वरं भस्मरुद्राक्षमाहात्यं सर्वकामसमर्थितं एतद्य शृणुयान्नित्यं माहात्यं परमं शुभं रुद्राक्षभस्मनोर्भक्त्या सर्वान् कामानवाप्नुयात् यः सर्वसुखं भुक्त्वा पुत्रपौत्रादि संयुतः लभेत् परत्र सन्मोक्षं शिवस्यादिप्रियो भवेत् विद्येश्वर संहितेयं कथिता वो मुनीश्वराः सर्वसिद्धिप्रदा नित्यं मुक्तिदा शिवशासनात् इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वर संहितायां साध्यसाधनखण्डे रुद्राक्षमाहात्यवर्णनं नाम पञ्चविंशोऽध्यायः समाप्तेयं प्रथमा विद्येश्वर संहिता। ओम इप्पो श्री शिवमहापुराणत்துல முதலாவது பகுதியான வித்யேஸ்வர சம்ஹித பூர்த்தியாச்சு 25 அத்தியாயங்கள். இனிமே அடுத்து நாம ஸ்ரீ சிவமகாபுராணத்துடைய இரண்டாவது பகுதி ருத்ர சம்ஹிதா, அது அடுத்து. ஓம்.